विद्याधीश गुरु। प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। वेदान्तसच्छास्त्रपुराणनिष्ठं वेदान्तिनं रामपदाब्जभङ्गं कारुण्यपूर्णं निजधर्मयुक्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। श्रीराघवेन्द्रं परितोषयन्तं श्रीशप्रियं सद्गुणशीलवन्तं तं पर्तगाळि सुयतिं गुणाढ्यं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। भूक्रोडभक्तं गुरुपुङ्गवन्तं स्मेराननं निर्मलशुद्धगात्रं विद्यार्थिसंसेव्यपदारविन्दं तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। श्रीरामनामामृतलेखयज्ञं गौडाख्यसारस्वतविप्रवर्यैः कृतं तु यत्प्रेरणया पवित्रं तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। गङ्गोत्रिदामोदरकुण्डयात्रा भक्त्या कृता येन मुकुन्दप्रीत्यै गङ्गोद्भवाङ्घ्रिं सततं नमन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। जीवोत्तमो योऽभिनवेति वित्तः ज्योतिष्यतन्त्रागमकोविदश्च जीवोत्तमानन्दकुलोद्वहन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। श्रीकृष्णनारायण वासुदेवं सम्पूर्णप्रज्ञं परिपूजयन्तं श्रीद्वारकानाथकराब्जजातं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। विद्याधिराजतीर्थानां स्तोत्रं सम्पत्प्रदायकं विनिर्मितं गिरीशेन मध्वमाधवभक्तिदम्। वेद वेदान्त। तर्कादि शास्त्रज्ञो यो निरोधनः। तं श्रीमदिन्दिराकान्ततीर्थं वन्दे तपोनिधिम्। ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ, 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 ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ, ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ, ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಹರಿ ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ. ಹರಿ ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ. ಭಕ್ತಿ ಇರಬೇಕು ಜ್ಞಾನಪೂರ್ವಕ, ಮುಕ್ತಿಯೇ ನಿಜ ಸುಖವೆಂಬೀ ತತ್ವವ ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ, ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ, ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ, ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ, ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ, ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ, ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ, ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ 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 ಯತಿವರರ ವಂದಿಸಿರೋ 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 ಯತಿವರರ. ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ, ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ, ಪಾಂಚಜನ್ಯಧರು ಪಾಂಡವ ಪಕ್ಷು ವೀರ ವಿಠಲ ಪತಗಾಳಿ, ವೀರ ವಿಠಲ ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ. विश्वव्यापको है विश्वाचे विप्रांक प्रियो, विश्वव्यापको है विश्वाचे विप्रांक प्रियो, विश्वकारणो विश्वरूपधरो, विश्वकारणो विश्वरूपधरो, ವಿಶ್ವನಾಥ ಪ್ರಿಯು ವಿಶ್ವಂಬರು ಹರಿ ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ. ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ, ಪಾಂಚಜನ್ಯಧರು ಪಾಂಡವ ಪಕ್ಷು ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ. भारी दयाळो करता भाविकांक सांभाळो शोक नाशको, भारी दयाळो करता भाविकांक सांभाळो शोक नाशको, तू सुखदायको भक्तांक सोणा, तू सुखदायको भक्तांक सोणा, दीनांचो नाथु श्री विठ्ठलो वीर विठ्ठला ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ. ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ, ಪಾಂಚಜನ್ಯಧರು ಪಾಂಡವ ಪಕ್ಷು ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ. ಜೀವೋತ್ತಮ ತೀರ್ಥಾಂಕ ಗೋಚರು ಜಲ್ಲ ಶಿಲಾನದೆ ತಟಾಂತೋ, ಜೀವೋತ್ತಮ ತೀರ್ಥಾಂಕ ಗೋಚರು ಜಲ್ಲ ಶಿಲಾನದೆ ತಟಾಂತೋ, ಯತಿವರ್ಯಾಂಕ ಸೇವೆ घेवचाक, ಯತಿವರ್ಯಾಂಕ ಸೇವೆ घेवचाक, ಪರ್ತಗಾಳಿ ತುರಪ್ಲೋ ಶ್ರೀಹರಿ ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ. ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ, ಪಾಂಚಜನ್ಯಧರು ಪಾಂಡವ ಪಕ್ಷು ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ ವೀರ ವಿಠಲ. ವಿಠಲ ವಿಠಲ ವಿಠಲ. विद्याधिराजतीर्थानां करकञ्जसमुद्भवं विद्याधीश गुरुं वन्दे मधुविद्या प्रवृद्धये मधुविद्या प्रवृद्धये. ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೆರೆವ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೆರೆವ ದಿವ್ಯ ಗುರುಗಳ ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ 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 ನಮೋ. ವಿದ್ಯಾಧಿರಾಜರ ಕರದಿಂದ ಕುಶಾವತಿ ನದಿ ತೀರದಲ್ಲಿ ಉದಯವಾದ ಜ್ಞಾನದ ಕಡಲು ವಿದ್ಯಾಧೀಶರ ಪಾದ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಪರಮ ಪಾವನ ದರ್ಶನದಿಂದ ಪರಮ ಪಾವನ ದರ್ಶನದಿಂದ ಕಾಯಲೆಮ್ಮನು ಅನವರತ ಕಾಯಲೆಮ್ಮನು ಅನವರತ ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ವಿದ್ಯಾಧೀಶರ ದಿವ್ಯ ಚರಣಕ್ಕೆ ನಮೋ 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 ನಮೋ. ರಾಮ ವಿಠಲ ಪಾದ ಕಮಲದಿ ರಂಗನಂದದಿ ಸದಾ ನಿರತ ಶಮದಮಾದಿಗಳ ಸಾಧನದಿಂದ ರಮಾವಲ್ಲಭನ ಭಕ್ತಿ ಪೂರ್ಣರ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಬಂದ ಕಳೆಯುವ. ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ, ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ, ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ, ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ. ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ, ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ, ವೈರಾಗ್ಯ ನಿಧಿಯ ಪರಮಹಂಸರ. ಆ ಹರಿಯ ಮಹಿಮೆಯ ತಿಳಿಸಲೆಂದು, ಸಕಲ ಸಜ್ಜನರ ಸಲಹಿರೆಂದು, ವಿಷ್ಣುದಾಸನು ಶರಣೆಂದು ಮಣಿದನು ಹರಿಗುರು ಚರಣ ಕಮಲಕ್ಕೆ. ನಮೋ ನಮೋ ಗುರುವರಿಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ನಮೋ ನಮೋ ಗುರುವರಿಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ನಿಮ್ಮ ಪಾದದ ದರುಶನದಿಂದ, ನಿಮ್ಮ ಪಾದದ ದರುಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ. ಬಂದ ಕಳೆಯೋ ಇಂದಿರಾಕಾಂತ, ಧಾರ್ಮಿಕ ಪದ ಕಮಲಾನಾಥ, ದಾರಿ ತೋರ ಕೊರಕಾನಾಥ, ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ, ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಬಂದ ಕಳೆಯೋ ಇಂದಿರಾಕಾಂತ, ಧಾರ್ಮಿಕ ಪದ ಕಮಲಾನಾಥ, ದಾರಿ ತೋರ ಕೊರಕಾನಾಥ. ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ, ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ, ಪರ್ತಗಾಣಿ ಜೀವೋತ್ತಮ ತೀರ್ಥ, ದ್ವಾರಕನಾಥ ತೀರ್ಥ, ವಿದ್ಯಾರಾಜ ತೀರ್ಥ. ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ, ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ. मनोजवं मारुतुल्यवेगं। ದಯಾನಿಧಿ ಭಕ್ತವತ್ಸಲ ಸೀತಾಪತಿ ರಾಮಚಂದ್ರ ವೀರವಿಠಲ ಮುಖ್ಯಪ್ರಾಣ ತಿಗಚರಣ ಸನ್ನಿಧಾನಾಂತು आयज दिसाक तिगचरण सन्निधानान समस्त गौर सारस्वत ब्रह्मवृंद तशीच आमगे शांतिकुंज श्रीवाश्रमाचे समस्त सदस्य अनेक आमी परमपूज्य स्वामी आज्ञा घेवन समस्त आमगे आयज दिसाचे महाविष्णू यजमान सर्व वेळ तुझ्या चरण सन्निधीचो प्रार्थना करून येतात। आमगे परमपूज्य विजयाधिराज तीर्थ स्वामील्या नावान हांगा चॅरिटेबल ट्रस्ट म्हणून आरंभ जावन 25 वर्सांनी हो एक रजत महोत्सवाचे संदर्भ अनेक परमपूज्य विद्याधीश स्वामीलो बी एक चातुर्मासाचे शुभ अवसर ह्या तरी परमपूज्य स्वाम्यांनी एक संकल्प म्हळ्यार एक धार्मिक प्रवृत्ती समाजांतून एक वृद्धी जावका, समाजांत एक संघटन जावका, बरे संस्कार संस्कृती जागृत जावका अशें म्हूण एक पण संकल्प केलो। त्याच प्रमाणाचेर समाज सन्मान मेळून एक प्रतिनित्य एक 4 दिवस पर्यंत स्वामी मार्गदर्शनाप्रमाणे यज्ञ आरंभ जालो। आज तिसरे दिवस हो तुझ्या चरण सन्निधानाची करता म्हणतो 11 यजमान तंग एक सेवा करचे बद्दल अथवा अनेक परमपूज्य स्वाम्या चातुर्मास स्वाम्याला आशीर्वाद मिळता आणि तुगेली बी एक सेवा करचे भूमिडी अवकाश अशें म्हणून मनाले कुंगेन सर्वांनी आज 11 यजमान हे माल प्रत्येकल्यान एक लघु विष्णू विधानाचे संकल्प करताय। तुगेल अनुग्रहान जयतन्य हांगा आयज दिवसाक लघु विष्णू विधान केले निमित्तान करता तंगेल कुटुंबान जीवनात उद्योग व्यवहारात घरांत शरीरात कसरे ते ತೊಂದರೆ ತಾಪತ್ರಯ ಕಷ್ಟ ದುಃಖ ಚಿಂತಾ दुस्वप्न दुष्यप्न दौर्मनस्य कसले दोषशील पक्षात हे पवमानाचे उद्घोषु आणि पवमानाचे हवन जाल्ले निमित्तान तुगेल पूर्ण प्रसन्नता प्राप्त जावका आणि सर्वदेव प्रीतिकरं विष्णोरेव विशेषतः तर पवमानाचे सर्व देवांक अत्यंत संतुष्टदायक यज्ञ हो जाल्यार परमात्मा तुका अनेक प्रीतीच्या यज्ञाविषयी तसलो हो म्हणून आपण सर्व आणि यजमानाने तुझ्या सन्निधानात हे लघु विष्णू विधान समर्पण केले निमित्तान तंगेल कौटुंबिक जीवनात तसेच सर्व आपत्ती विपत्तीतून परिहार केले जावका। मुख्य म्हळ्यार कसले काया वाचा मनसा ज्ञानान अज्ञानान प्रमादान कसले पाप केलेले पक्षात पाप निर्वहणे तुझ्या तर ते पवमानाचे एक उपासना केले म्हणून जाल्यार सर्व पाप निवारण जावन पुण्यफल प्राप्तता अशें म्हणून ते पवमान कल्पान सांगितलें आसा। तसलें ते सर्व श्रुती स्मृती पुराण वक्त फल समांग समस्त यजमान वर्गाक प्राप्त जावका आणि तांकां उद्योग व्यवहार आनीक वैदिक वृत्ती कोणी आसत मुंबईत म्हणून आपल्याला तांगेले वैदिक वृत्तींचो तांणी निष्ठेन सर्व कर्तव्य यजमान वर्गाचे भितून ते धार्मिक कर्तव्य केले निमित्तान यजमान वर्गाक बी समाधान जावका संतुष्ट जावका आणि हांणी हांगेल उपासना केली तसो देवा उगास कोर यजमानान दिलेला आशीर्वाद तो बी फलप्रद जाम यजमान पुरोहिताले संस्कृती संस्कार आणि तसले एक संघटना परस्परान प्रेम प्रीती विश्वास बरे रीतीन घडोवन दिवचो तशी जे वै वृत्ती उद्योग व्यवहार करून आशिल्ली बी यजमान आसय म्हणून आपले तांगेली बी वृत्ती क्षेत्रा भितर तुझं पूर्ण कृपादृष्टी जावन घेवन आजपर्यंत स्वाम्याली समाजाची गुरु सेवा देवसेवा करून समस्त कुटुंबात सर्वांक आयुष्य आरोग्य सुख सौभाग्य अनुग्रह कर सर्व तांगेले मनोभेट सिद्धी कर। आयज दिवसा तुज्या सन्निधानान संकल्प केल्ले लघु विष्णू विधान परमपूज्य स्वाम्याला आशीर्वादान तुगेल अनुग्रहान आमकां सर्व कुटुंबाक बरें घडलें बरें जालें म्हणली ही कीर्ती घेवन सर्व रितीन रक्षण करून बरेपण करतलो तुजे देवा वीर विठ्ठला सीता रामचंद्रा मुख्य प्राणा अनुग्रह कर रक्षण कर बरें। एक नमस्कार करा प्रदक्षिण करा। यजामदेवान्यदेशक्रमावमाध्याय शस्यं स्वावृक्षदेवाः नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। श्रीरामनामामृतलेखयज्ञं गौडाख्यसारस्वतविप्रवर्यैः कृतं तु यत्प्रेरणया पवित्रं तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। गंगोत्री दामोदर कुण्डयात्रा भक्त्या कृता येन मुकुन्द प्रीत्यै गंगोद्भवाङ्घ्रिं सततं नमन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। जीवोत्तमो योऽभिनवेति वित्तः ज्योतिष्यतन्त्रागमकोविदश्च जीवोत्तमानन्दकुलोद्वहन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। श्रीकृष्णनारायण वासुदेवं सम्पूर्णप्रज्ञं परिपूजयन्तं श्रीद्वारकानाथकराब्जजातं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। विद्याधिराजतीर्थानां स्तोत्रं सम्पत्प्रदायकं विनिर्मितं गिरीशेन मध्वमाधवभक्तिदम्। वेद वेदांत तर्कादि शास्त्रज्ञो यो निरोधनः तं श्रीमदिन्दिराकान्ततीर्थं वन्दे तपोनिधिम्। ವಂದಿಸಿರೋ ಯತಿವರರ ವಂದಿಸಿರೋ ಯತಿವರರ ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ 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 ಯತಿವರರ ವಂದಿಸಿರೋ ಯತಿವರರ. ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ. ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ. ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ, ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಹರಿ ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ. ಹರಿ ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ. ಭಕ್ತಿ ಇರಬೇಕು ಜ್ಞಾನಪೂರ್ವಕ ಮುಕ್ತಿಯೇ ನಿಜ ಸುಖವೆಂಬೀ ತತ್ವವ ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ, ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ, ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ. ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ. ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ, ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ, ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ, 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 ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ, ವಂದಿಸಿರೋ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ, ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ, ಪಾಂಚಜನ್ಯಧರು ಪಾಂಡವ ಪಕ್ಷು ವೀರ ವಿಠಲ ಪತಗಾಳಿ, ವೀರ ವಿಠಲ, ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ, ವೀರ ವಿಠಲ. ವಿಶ್ವ विश्वव्यापको है विश्वाचे विप्रांक प्रियो। विश्वव्यापको है विश्वाचे विप्रांक प्रियो। विश्वकारणो विश्वरूपाधरू। विश्वकारणो विश्वरूपाधरू। विश्वनाथ प्रियो विश्वंभरु हरि वीर विठ्ठला पर्तगाळि वीर विठ्ठला। कुंडलीक प्रिय पावन मूर्ती पांचजन्यधरु पांडव पक्षु वीर विठ्ठला पर्तगाळि वीर विठ्ठला। भारी दयाळो करता भाविकांक सांभाळो शोक नाशको। भारी दयाळो करता भाविकांक सांभाळो शोक नाशको। तू सुखदायक भक्तांक सोणा। तू सुखदायक भक्तांक सोणा। दीनांचो नाथ श्री विठ्ठलो वीर विठ्ठला पर्तगाळि वीर विठ्ठला। कुंडलीक प्रिय पावन मूर्ती पांचजन्यधरु पांडव पक्षु वीर विठ्ठला पर्तगाळि वीर विठ्ठला। जीवोत्तम तीर्थांक गोचरु जल्लो शिलानदे तटांतो। जीवोत्तम तीर्थांक गोचरु जल्लो शिलानदे तटांतो। यतिवर्यांक सेवे घेवचाक। यतिवर्यांक सेवे घेवचाक। पर्तगाळी तुरपलो श्री हरी वीर विठ्ठला पर्तगाळी वीर विठ्ठला। वीर विठ्ठला पर्तगाळी वीर विठ्ठला। कुंडलीक प्रिय पावन मूर्ती पांचजन्यधरु पांडव पक्षु वीर विठ्ठला पर्तगाळि वीर विठ्ठला। वीर विठ्ठला विठ्ठला विठ्ठला। विद्याधिराजतीर्थानां करकञ्जसमुद्भवम् विद्याधीश गुरुं वन्दे मधुविद्या प्रवृद्धये मधुविद्या प्रवृद्धये। विद्याधिराज बुद्धि विद्याधीशा। नमो नमो ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ. ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಬಂದ ಕಳೆಯೊಳಿ ನಿರಾಕಾಂತ ಕಾಮಿತ ಫಲ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ಪರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೆರೆವ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೆರೆವ ದಿವ್ಯ ಗುರುಗಳ ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ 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 ನಮೋ. ವಿದ್ಯಾಧಿರಾಜರ ಕರದಿಂದ ಕುಶಾವತಿ ನದಿ ತೀರದಲ್ಲಿ ಉದಯವಾದ ಜ್ಞಾನದ ಕಡಲು ವಿದ್ಯಾಧೀಶರ ಪಾದ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಬಂದ ಕಳೆಯೊಳಿ ನಿರಾಕಾಂತ ಕಾಮಿತ ಫಲ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ಪರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಪರಮ ಪಾವನ ದರ್ಶನದಿಂದ ಪರಮ ಪಾವನ ದರ್ಶನದಿಂದ ಕಾಯಲೆಮ್ಮನು ಅನವರತ ಕಾಯಲೆಮ್ಮನು ಅನವರತ ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ವಿದ್ಯಾಧೀಶರ ದಿವ್ಯ ಚರಣಕ್ಕೆ ನಮೋ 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 ನಮೋ. ರಾಮ ವಿಠಲ ಪಾದ ಕಮಲದಿ ರಂಗನಂದದಿ ಸದಾ ನಿರತ ಶಮದಮಾದಿಗಳ ಸಾಧನದಿಂದ ರಮಾವಲ್ಲಭನ ಭಕ್ತಿ ಪೂರ್ಣರ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಬಂದ ಕಳೆಯೊಳಿ ನಿರಾಕಾಂತ ಕಾಮಿತ ಫಲ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ಪರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ವೈರಾಗ್ಯ ನಿಧಿಯ ಪರಮಹಂಸರ ಆ ಹರಿಯ ಮಹಿಮೆಯ ತಿಳಿಸಲೆಂದು ಸಕಲ ಸಜ್ಜನರ ಸಲಹಿರೆಂದು ವಿಷ್ಣುದಾಸನು ಶರಣೆಂದು ಮಣಿದನು ಹರಿಗುರು ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ. ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ, ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ. ಬಂದ ಕಳೆಯೋ ಇಂದಿರಾಕಾಂತ ಕಾಮಿತ ಪ್ರದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಬಂದ ಕಳೆಯೋ ಇಂದಿರಾಕಾಂತ ಕಾಮಿತ ಪ್ರದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश पर्तगाणि जीवोत्तम तीर्थ द्वारकनाथ तीर्थ विद्याधिराज तीर्थ जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश। पद्मनाभाले शिष्य इंदिरा तीर्थ महामुनिवर श्री कमलनाथ तीर्थ पद्मनाभाले शिष्य इंदिरा तीर्थ महामुनिवर श्री कमलनाथ तीर्थ कमलनाथाले शिष्य द्वारका तीर्थ द्वारकनाथांगेले विद्याधिराज तीर्थ जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश। कांताले ग्रंथ भारी सुंदर द्वैत मंडन आणि द्वैतार्थ मंजरी इंदिरा कांताले ग्रंथ भारी सुंदर द्वैत मंडन आणि द्वैतार्थ मंजरी संस्कृत साहित्य उत्तम पंडित संस्कृत साहित्य उत्तम पंडित शिष्य जनांगेले प्रेम अखंडित शिष्य जनांगेले प्रेम अखंडित जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश। एक नंबर कोण मानतो? सुदामानंद भटमाम एक नंबर, 2 नंबर अनंत सुदाम भट, नंबर 3 त्रिविक्रम माधव आचार्य त्याच्या 3 नंबरावर बसतात यजमान। चौथे कुंडा भितर वेदमूर्ती गोविंद आचार्य, पांचव्या कुंडा भितर वेदमूर्ती वेंकटेश माधव भट लास्ट पांचव्या कुंडात। सट्टे कुंडा भितर येते वैरी रवींद्र मोहनदास आचार्य हंगा। सातव्या कुंडान भितर रामकृष्ण वेंकटेश भट, आठव्या कुंडान भितर श्रीनिवास सावळा भट, गोविंद सावळा भट, संजय तो तसा नाही मिळणार, तो या बाजूने वेगळ्या अँगलने। कमी पडले दुसरा साईज एक मिनिट थांबा, एक मिनिट काय घेतलं? थांबा थांबा थांबा, एक मिनिट बॅलन्स नाही क्रॉस झालं। श्रीद्वारकानाथ कराब्जजातं विद्याधिराजं शरणं प्रपद्ये, विद्याधिराजं शरणं प्रपद्ये। विद्याधिराजतीर्थानां स्तोत्रं संपत्प्रदायकं विनिर्मितं गिरीशेन मध्वमाधव भक्तिदम्। वेद वेदांत तर्कादि शास्त्रज्ञो यो निरोधनः तं श्रीमदिन्दिराकान्ततीर्थं वन्दे तपोनिधिम्। ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ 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 ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ, ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ, ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. सर्व तुम्ही वैदिक वृत्ती करतलेचे आणि वैदिक धार्मिक विधान कसं नाही म्हणल्यार तुमकां अनेकले मार्गदर्शन कसं त्या गेल्या ना. आज हांव विशेष कसं भाशण करते बसना. मुख्य म्हळ्यार पयले हांव मोबायल पयले बगलेन दवरता. मोबायल हे काळ खंय योग्य जागेर दवरता पळया, ताके जागेर योग्य जागेर दवरा, नाल्यार सायलंट करून दवरा. बाकी पुन्हा काम कार्य पहिले सुमार भाषण केलं म्हणजे पैसे सांगायचे. आज पुन्हा कुठं कसली कोण विशेष सांगा म्हणून संकल्प आंदोलन पुन्हा करतले. तो एक मान्य म्हणजे सांगते. आता हे एक महाविष्णू पवमान कसल की म्हळ्यार ऋग्वेदांतुले 10,000 भितरी अत्यंत श्रेष्ठतम मंत्र. इमे मंत्राः श्रेष्ठाः कामदुघाः सुधा स्यन्दिनश्च. ಇಮೇ ಮಂತ್ರಾಃ 10,000 ಮಂತ್ರಗಳಲ್ಲಿ 610 ಮಂತ್ರ ಅತ್ಯಂತ ಶ್ರೇಷ್ಠತಮ. ಪರಮಾತ್ಮ ಸರ್ವದೇವ ಪ್ರೀತಿಕರಂ ವಿಷ್ಣೋರೇವ ವಿಶೇಷತಃ ಸರ್ವದೇವಾಂಗ ವಿಷ್ಣು ಪರಮಾತ್ಮ ಅತ್ಯಂತ ಖುಷಿ ದೇವಾದ ಪರಮಾತ್ಮ ಪವಮಾನ ಭಾರಿ ಸಂತೋಷ तो अनिक कामदुघाः हे मंत्र मनात ही इच्छा शीघ्रातिशीघ्र सत्य जावं ते आमगेले संकल्प सिद्ध सुधा सिद्धिनश्च अमृत तितलें आयुष्य आरोग्य सामर्थ्य देहांत तेज हे सर्व पवमान हवनान मनुष्याक प्राप्त जाता. आनीक सर्वदेव प्रीतिकरं परमात्मा अत्यंत लागींच मंत्र म्हळ्यार आमी हट परमात्मा हे मंत्र खंयची खंयची चित्रां दाखयताची अथवा मोबायल दाखयताची मोबायल हातान दिले चेडूं सांगता म्हूण ना सांजो अभ्यास करून आजून काम ना जाल्यार हें तशें तशी ते मंत्रान पयलीं चेडवांक खावो खायले जेवो खायले हट केले तरी तांकां सांगून तांकां चेडवांक उंचानो जेवो जें खावचें म्हणा फुडें कशी ते आमी उत्सवा भितर कशी तांकां तांगेले खुशयेचे उलोवप भितर ती चेडूं खुशी जावन अशी आहार स्विकार करता की तशी हे पवमान मंत्राचें हवन केलें म्हणजें हे मंत्राचे उद्घोष अथवा हे मंत्र ऐकले म्हणजें मनुष्याले जन्म जन्मांतरांतील सर्व पाप परिहार अनेक हरे राम हरे पापम परमात्माने स्मरण केलेल्या विष्णु परमात्मा पाप निर्वहणे हरिनाम स्मरण अथवा वेद मंत्राचे पठन हे पाप परिहार खातीर परमात्मा काम पाप परिहार करचे म्हणा फुडें उपासना आजी महाविष्णु हे 11 कुंडा महाविष्णु महायज्ञ प्रत्येकले तुम्ही प्रत्येकले एक लघु विष्णु सेवादार जावन आजी पुरा सेवा करचे काम बशिले आसे म्हणा फुडें आजी परम पूज्य स्वाम्याले उपस्थितींतु हो महाविष्णु यज्ञ संपूर्ण जग तसलो संदर्भ तुमकां तुम्ही संपादन केलेले धनांतो योग्य विनियोग करचे व्हड एक अवकाश दिल्लो आसा म्हणा फुडें सर्व ब्राह्मणत्वाक संरक्षणे ब्राह्मणाचे वैदिक अवश्य जावचें आसा आज लघु कोण परिहार केले जायना प्रतिनित्य होमान करतले होमान कोरून आमगेले वैदिक वृत्तीचे एक साकार यजमानाचे आशीर्वाद तो समस्त फलप्रद जावंक जाय एक आत्मबल आत्मतेज असल ते परमात्मा अनुग्रह प्राप्त जावचे यजमानाचे दिलेले आशीर्वाद तो फलप्रद जाता अनेक सर्व मनोभीष्ट सिद्धी जाता आता पुरा यजमान अनेक सूर करया। पठनाभिषेकाच्च हवनादिष्टसिद्धिदं तर पवमानाचे पठन केले निमित्तान आणि अभिषेक केले म्हणजे एक पठन नाही अभिषेक तर हवन हवना इष्टसिद्धिदं हवना केले यत्न केले म्हणजे ते पवमान मंत्रान यत्न केलो ते निमित्तान मनुष्यान कसल संकल्प केले कार्य सर्व ते कार्य तो महाविष्णु फलप्रद करेशिता फलप्रद जाता आणि मनुष्याक धार्मिक प्रवृत्ती अभिवृद्धी करता आणि आम्ही केलेले सर्व काया वाचा मनसा सर्व पाप निवृत्तीचो मार्ग हे पवमानान आमकां मेळतलें। सुरू करूया तुमगेले यजमान बरं तुमगेले लागी बसले बे हा पांय पडा तुमगेले कुलदेवार आनी उडगास करा स्वाम्याल उडगास करा हांव बी सर्व तुमकां वैदिका नमस्कार करून घेनो कार्य आरंभ करता। सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो गुरुभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः विजयाय नमः पद्मनाभाय नमः नारायणाय नमः शङ्करणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ राघवाय नमः ॐ जयराय नमः ॐ हरये नमः ॐ श्रीकृष्णाय नमः पुनराजभ्यो ॐ श्रीकेशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ शङ्करणाय नमः ॐ वासुदेवाय नमः ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ धनाय नमः ॐ वेदाय नमः ॐ हरे नमः ॐ श्रीकृष्णाय नमः। पवित्रं धृत्वा पवित्रं ते विततं ब्रह्मणस्पदे प्रभुर्गात्राणि पर्येषि विश्वताः अत अप्ततनूर्न तदामो अश्नुते श्रुतासैद्वहं तत्सत्समाशता पवित्रं धृत्वा प्रणवस्य परमेष्ठि परब्रह्मर्षि परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः। ॐ भूः ॐ भुवः ॐ स्वाहा ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। आपो ज्योतिरसोमृतं ब्रह्म भूर्भुवस्वरोम्। प्रथम जावन गणपती पूज धोरणो कार्यक्रम आरंभ जाता। महागणपतीन स्मरण करा। ओम सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लंबोदरश्च विकटो विघ्ननाशो गणाधिपः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वारशैतानि नामानि यः पठे शृणुयादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। लक्ष्मीनारायणं वन्दे तद्भक्तः प्रवरो हि यः श्रीमदानन्दतीर्थाख्यं गुरुस्तञ्च नमाम्यहम्। वेदे रामायणे चैव पुराणे भारते तथा आदावन्ते च मध्ये च विष्णुः सर्वत्र गीयते। सर्वविघ्नप्रशमनं सर्वसिद्धिकरं परं सर्वजीवप्रणेतारं वन्दे विजयदं हरिम्। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् एषां हृदिस्थो भगवान् मङ्गलाय तनो हरिः। तदेव लग्नं धुजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते गृहं स्मरामि। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानेतिर्मतिर्मम। सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वराः देवादिशन्तु नः सिद्धिं ब्रह्मेशान जनार्दनाः। पायं श्री लक्ष्मीनारायणाभ्यां नमः, ब्रह्मा सरस्वतीभ्यां नमः, वायुभारतीभ्यां नमः, उमामहेश्वराभ्यां नमः, शचीपुरन्दराभ्यां नमः, मातापितृभ्यो नमः, इष्टदेवताभ्यो नमः, कुलदेवताभ्यो नमः, ग्रामदेवताभ्यो नमः, स्थानदेवताभ्यो नमः, वास्तुदेवताभ्यो नमः, आदित्यादिनवग्रहदेवताभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो गुरुभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। मणा उट्टुलोक यजमान प्रारंभ कार्यं निर्विघ्नम् अस्तु इति भवन्तो ब्रुवन्तु। प्रारंभ कार्यं निर्विघ्नमस्तु शुभं शोभनम् अस्तु इति भवन्तो ब्रुवन्तु। शुभं शोभनमस्तु। न जाने कर्म यत्किञ्चिन्नापि वैदिकलौकिके न निषेधविदर्विष्णुं तवदासोऽस्मि केवलं ब्रह्मान्ता गुरवः साक्षादिष्टं दैवं श्रीहपतिः आचार्या श्रीमदाचार्या सन्तु मे जन्म जन्मनि। श्रीरामकृष्ण गोविन्द गोविन्द श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमाने अध्यात्मन् ब्रह्माण्डे भूर्लोके जम्बुद्वीपे भरतखण्डे भारतवर्षे श्रीपरशुरामक्षेत्रे सह्यावर्ते नैमिषारण्ये दण्डकारण्ये गौतमाश्रमे गोदावर्याः दक्षिणे तीरे ब्रह्मणोऽस्य द्वितीय परार्धे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगचतुष्के अत्र कलियुगे प्रथमचरणे बौद्धावतारे श्रीशालिवाहनशके वर्तमाने शोभकृत्नाम संवत्सरे दक्षिणायणे वर्षरतौ निज श्रावणमासे शुक्लपक्षे अद्य तृतीयायां तिथौ अद्य वासरः स्थिरवासरयुक्तायां विष्णुनक्षत्रे विष्णुयोगे विष्णुकरणे एवं गुणविशेषेण विशिष्टायां शुभपुण्यतिथौ श्रीमन्मध्वाचार्याणां हृत्कमलमध्ये निवासी अनंतकल्याण गुणपरिपूर्ण क्षीराब्धिशायी श्रीमद्वल्लभ श्रीविष्णु प्रेरणया श्रीविष्णु प्रीत्यर्थम। तुम्ही गोत्र नक्षत्र राशी सांगा भट मला। एवं उट्टुलोक म्हणा यजमान। हां, एवं मम कुटुंबीयानां आबाल वृद्ध स्त्री पुरुषाणां जन्मकुंडल्यां। गोचरी मार्गेण चतुर्थ अष्टम द्वादश राशिषु स्थितानाम् आदित्य चंद्र अंगारक बुध बृहस्पति शुक्र शनैश्चर राहु केतु एतेषां नवानां ग्रहाणां सद्यः प्रचलित दशा भुक्ति निमित्तेन जनित समस्त आध्यात्मिक आधिदैविक आदिभौतिक तापत्रय अथवा समस्त ग्रहपीडा निवारण अर्थं तथा च मे गर्भे वसतः जातस्य जायमानस्य वर्धमानस्य च यदुग्रं पापं मातृ पितृ वचन उल्लंघनात् स्थावर जंगम हरणात् गोवधात् चौर्यात् स्त्री वध आचरणात् क्रयविक्रयात् योनिदोषात् अभक्ष्य भक्षणात् अभोज्य भोजनात् असत् प्रतिग्रहात् असंभोजनाच्च यत्किल्बिषं ब्रह्महत्या सुरापान स्वर्णस्तेय वृषलिगमन मैथुन संगम गुरुदार गमनाच्च यत्पापं तत् पाप प्रशमन अर्थम अज्ञानाच्च यत्पापम् अयाच्य याचनात् अयाज्य याजनात् अमंत्रम् अन्न भोजनाच्च यत्पापम् औपासन वैश्वदेव अकरणाच्च यत्पापं कृत नित्य संध्यावंदन गायत्री जप लोप जनित उत्पादित यत पापं तत्पाप क्षय पूर्वकं जन्मनः सकाशात् अद्य यावत्काल पर्यन्तं कृत अनेकानेक कायिक वाचिक मानसिक सांसर्गिक ज्ञात अज्ञात रहसि प्रकाशे कृतानां संवत्सर कृत अशेष पाप क्षयद्वारा पापापहर्ता श्री महाविष्णोः परम अनुग्रह प्राप्त्यर्थं नियतम् अस्माकं सर्वेषां सहकुटुम्बानां क्षेम स्थैर्य विजय अभय अभ्युदय आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थं तथा च सकल अपमृत्यु ध्रुवमृत्यु आदि सप्तविध मृत्युपीडा परिहार अर्थं श्री हरिवायु अनुग्रहेण अखंड आयुः देहे उत्तम आरोग्य स्थिरता वज्रवत दृढ़कायता सिद्ध्यर्थं ज्ञान भक्ति वैराग्य सिद्ध्यर्थं श्री मध्वांतर्गत श्री मुख्यप्राण अंतर्गत श्री महाविष्णु कृपानुग्रहेण चिंतित समस्त सन्मनोरथ सिद्ध्यर्थं समस्त सन्मंगल प्राप्त्यर्थं अद्य श्री भारतीश मुख्यप्राण अंतर्गत सीतापति रामचंद्र वीरविठ्ठल सन्निधौ लघुविष्णु जपहोम विधानम् अहम् आचार्यादि ब्राह्मण सहाय्येन अहं करिष्ये। यजमानेल्या उदागाल म्हणून सांगा। तदंग तदुक्त देवता आवाहन स्थापन तत्पूजनं च करिष्ये। होमं कर्तुं स्थण्डिलोल्लेखनाद्यग्नि प्रतिष्ठापन विहित हवनाख्यं कर्म करिष्ये। तदंगतया आदौ शुद्ध्यर्थं वृद्ध्यर्थम् अभ्यायुष्कामावाप्त्यर्थं ब्राह्मणे सह स्वस्ति पुण्याह वाचनाख्यं कर्म करिष्ये। एतत् सकलकार्य निर्विघ्नता सिद्ध्यर्थं महागणपति पूजनं च करिष्ये। जपहोमादि कर्म कर्तुम् आचार्यादिरत्विवर्णं करिष्ये। पहिलं गणपती स्मरण करून निर्विघ्नान कार्य जावबद्दल आरंभत। ओम भूः गणपतिं आवाहयामि भुवः गणपतिं आवाहयामि स्वः गणपतिं आवाहयामि भूर्भुवः गणपतिं आवाहयामि। गणानां त्वा शौनको गणपतिर्जयति गणपत्यावाहने विनियोगः। ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोतिभिः सीदसादनं ऋद्धिबुद्धिसहितं गणपतिं साङ्गं सपरिवारं सायुधं सशक्तिकमत्र आवाहयामि स्थापयामि पूजयामि नमः। भो गणपते अत्रागच्छ ह्य तिष्ठ पूजां ग्रहणवरदो भव। ओम भूर्भुवस्वर महागणपतये नमः ध्यायामि। ओम भूर्भुवस्वर महागणपतये नमः आवाहयामि। महागणपतये नमः आसनार्थे अक्षतान् समर्पयामि। ओम भूर्भुवस्वर महागणपतये नमः पादयोः पाद्यं समर्पयामि। ओम भूर्भुवस्वर महागणपतये नमः हस्तयोः अर्घ्यं समर्पयामि। ओम भूर्भुवस्वर महागणपतये नमः केशवाय नमः नारायणाय नमः माधवाय नमः आचमनं समर्पयामि। ओम देवस्य त्वा सवितुः प्रसवेश्वनोर्बाहुभ्यां पूष्णो हस्ताभ्यां महागणपतये नमः स्नानं समर्पयामि। ओम भूर्भुवस्वर महागणपतये नमः वस्त्रोपवस्त्रार्थे अक्षतान् समर्पयामि। ओम भूर्भुवस्वर महागणपतये नमः उपवीतार्थे अक्षतान् समर्पयामि। ओम भूर्भुवस्वर महागणपतये नमः विलेपनार्थे श्रीगन्धं समर्पयामि। ऋद्धिबुद्धिभ्यां नमः हरिद्रां समर्पयामि कुङ्कुमं समर्पयामि। ओम भूर्भुवस्वर महागणपतये नमः अलङ्कारार्थे दूर्वाङ्कुरान् समर्पयामि। ओम भूर्भुवस्वर महागणपतये नमः माल्यार्थे पुष्पं समर्पयामि। ओम वनस्पत्युद्भो धूपो गन्धाढ्यो गन्धोत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। ओम महागणपतये नमः धूपमाघ्रापयामि। साज्यन्त्रिवृत्तसंयुक्तं वह्निना योजितं मया दीपं ग्रहाण देवेश त्रैलोक्यतिमिरापह भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाद्घोरा दीपज्योतिर्नमोऽस्तु ते। महागणपतये नमः धूपं समर्पयामि दीपं समर्पयामि। नैवेद्यार्थे स्थापितकदलीफलताम्बूलनैवेद्यं निवेदयामि। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं त्वर्तेन बर्हिञ्जामि अमृतोपसरणमसि। ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा। नैवेद्यं समर्पयामि। नैवेद्यमध्ये पानीयम् उत्तरापोषणमस्तप्रक्षारणं मुखप्रक्षारणं करोद्वर्तनार्थे चन्दनं मुखवासार्थे पूगीफलताम्बूलं पूजाषाड्गुण्यार्थं हिरण्यपुष्पदक्षिणां समर्पयामि। ॐ श्रिये जातश्रिय आनिरीयाय श्रियं वयो जरितृभ्यो ददाति श्रियं वसानामृतत्वमायन भवन्ति सत्या समिधामितद्रौ श्रिय एवैनन्तच्छ्रियामां ददाति सन्ततमृचावहट्कृत्यं सन्तत्ये सन्धीयते प्रजया पशुभिर्य एवं वेद। ॐ भूर्भुवस्वर महागणपतये नमः मङ्गलनीराजनं समर्पयामि। पवित्र काण आरती घेया। आरती घेऊन झाल्यानंतर हात धुवून घेया। ओम निषुसीद गणपते गणेषु त्वामाहुर्विप्रतमङ्गवीनां नर्हृते त्वत्क्रियते किञ्चनारे महामर्कं मोघवं चित्रमर्चा। महागणपतये महामंत्रपुष्पांजलिं समर्पयामि। पाय पडा। महागणपतीला स्मरण करून कसले विघ्न असले परिहार करा म्हणून सांग गणपतीला प्रार्थना करून घ्या। म्हणा वक्रतुंड महाकाय कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा प्रार्थनां समर्पयामि। अनेन संकल्पितकार्यनिर्विघ्नता सिद्ध्यर्थं महागणपतिपूजनेन भगवान् महागणपत्यन्तर्गत विश्वंभर प्रियतां तत्सत् श्रीकृष्णार्पणमस्तु। यस्य वाक्यं सर्वह्रियाते नोच्यते सा देवता यदक्षरपरिमाणं तच्छन्दः। भूप्रार्थनादो विनियोगः। ॐ महिद्यौ पृथिवी च नैमयद्यमिमिग्धां बिभ्रतां नो भ्रीमभिः ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै कृणोति ब्राह्मणत्वं राजन् पारयामसि। ॐ आकलशे गुधावति पवित्रे परिहुच्यते उक्थैर्यज्ञेषु वर्धते इमं मे गङ्गे यमुने सरस्वती शुतो द्रस्तोमं सजतापरुण्या असिग्नियामरुद्रदेवितस्तयार्जिकीये शृणुया व्योमया। ॐ गन्धद्वारां दुराधर्गां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियम्। ॐ काण्डात् काण्डात् प्ररोहन्ति परुषः परुषः परे एवानो दूर्वे प्रतनो सहस्रेण च तेन च। ॐ अश्वत्थेवो निषदनं व्रणेवो सरिकृता गोभाजयत् किलातयत्सन्वथ पुरुषम्। ॐ या फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वं हसः। ॐ सहि रत्नानि दाशुषे स्वाति सविता भगाः तं भागं चित्रमीमहे। हिरण्यरूपस्य हिरण्यसन्दृग्बार्वात्सेदु हिरण्यवर्णः हिरण्ययात्परि हिरण्यदादत्यन्नमस्मै। ॐ युवासु आसा परिवीता आगात्सौ श्रेयान् भवति जायमानः तन्धीरास कवय उन्नयन्ति स्वाद्यो मनसा देवयन्ताः पूर्णादर्विपरापरत्पूर्णा पुरापता वस्नेव विक्रीणावः शमुर्जं शतक्रतो। ॐ भूः वरुणम् आवाहयामि भुवः वरुणम् आवाहयामि स्वः वरुणम् आवाहयामि भूर्भुवः स्वः वरुणम् आवाहयामि तत्त्वायामि शनोष्ये पूर्णत्रुटुप उत्तरकलशे वरुणावाहनि विनियोगः। ॐ तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्तेजमानो हिर्भिः अहेळमानूर्णेह बुद्धिरोगं समानायुः प्रमुखीः कलशे वरुणं साङ्गं सपरिवारं सायुधं सशक्तिकमत्र आवाहयामि स्थापयामि पूजयामि नमः। भो वरुण अत्रागच्छ इह तिष्ठ पूजां ग्रहाणवरदो भव वरुणाय नमः ध्यायामि। ॐ भूर्वस्वरवरुणाय नमः। श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं समनोहरं विलेपनं सुरश्रेष्ठ प्रीत्यर्थं प्रतिगृह्यतां गन्धं समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यतां पुष्पं समर्पयामि। वरुणपत्नीभ्यां नमः। हरिद्रां कुङ्कुमं समर्पयामि। ॐ वनस्पत्युद्भवो धूपो गन्धाढ्यो गन्ध उत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाग्रापयामि। ॐ साज्यं त्रिवर्तसंयुक्तं वह्निना योजितं मया दीपं ग्रहाण देवेश त्रैलोक्यतिमिरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाद्घोरा दीपज्योतिर्नमोऽस्तु ते। वरुणाय नमः। धूपदीपं समर्पयामि। नैवेद्यार्थे स्थापितकदलीफलताम्बूलनैवेद्यं निवेदयामि। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं त्वर्तेन परियुञ्जामि अमृतोपसरणमसि। ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा। नैवेद्यं समर्पयामि। नैवेद्यमध्ये पानीयम् उत्तरापोषणं हस्तप्रक्षालनं मुखप्रक्षालनं करोद्वर्तनार्थे चन्दनं मुखवासार्थे पूगीफलताम्बूलं हिरण्यपुष्पदक्षिणां समर्पयामि। ॐ श्रिये जात श्रिय निरीयाय श्रियं वयोजरितृभ्यो ददाति श्रियं वसानामृतत्वमायन् भवन्ति सत्यासमिथामि तद्रौ श्रिय एव एनन्तच्छ्रियामा ददाति सन्ततमृचावषट्कृत्यं सन्तत्यै सन्धीयते प्रजया पशुभिर्य एवं वेद। ॐ भूर्भुवस्वरवरुणाय नमः। मंगलनीराजनं समर्पयामि। पवित्र काण आरती घ्या। आरती घेऊन झाल्यानंतर हात धुवून घ्या। ॐ उदुत्तमं मुमुग्धिनो विपाशं मध्यमं चृता अवाधमानि जीवसे। वरुणाय नमः। मन्त्रपुष्पाञ्जलिं समर्पयामि। नमस्करोमि। पाशपाणि नमस्तुभ्यं पद्मनि जीवनायक पूजावसानपर्यन्तं तावत् त्वं सुस्थिरो भव। वरुणाय नमः। प्रार्थनां समर्पयामि। अनेन वरुणपूजाराधनेन जलदेवता महावरुणः प्रीयतां प्रीतो भवतु तत्सत् श्रीकृष्णार्पणमस्तु। कलशाराध्य। ॐ कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः। अत्र गायत्री सावित्री शान्तिः पुष्टिकरी तथा आयान्तु मम मणा शान्त्यर्थं दुरितक्षयकारकाः सर्वे समुद्राश्रितस्तीर्थानि जलदानदाः आयान्तु यजमानस्य दुरितक्षयकारकाः। उत्तरकलशे अक्षतान् निक्षिपेत। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो गुरुभ्यो नमः। ब्राह्मणेभ्यो नमो नमः। अवनिकृत जानुमण्डलः कमलमुकुलसदृशमञ्जनं चिरस्याधाय दक्षिणेन पाणिना सुवर्णपूर्णकलशं धारयित्वा आशिषः प्रार्थयते प्रार्थनामाह। एताः सत्याः आशिषः सन्तु दीर्घा नागा नद्यो गिरयः। त्रीणि विष्णुपदानि च तेनायुः प्रमाणेन पुण्याहं दीर्घमायुरस्तु पुण्याहं दीर्घमायुरस्तु पुण्याहं दीर्घमायुरस्तु। ब्राह्मणहस्ते शिवा आपः सन्तो सन्तु शिवा आपः सौमनस्यमस्तु अक्षतञ्चारिष्टञ्चास्तु गन्धाः पान्तु सौमङ्गल्यञ्चास्तु अक्षताः पान्तु आयुष्यमस्तु पुष्पाणि पान्तु सौश्रियमस्तु ताम्बूलानि पान्तु ऐश्वर्यमस्तु दक्षिणाः पान्तु बहुदेयञ्चास्तु दीर्घमायुश्रेयशान्तिः पुष्टिस्तुष्टिश्चास्तु श्रीर्यशो विद्या विनयो वित्तं बहुपुत्रञ्चायुष्यञ्चास्तु यं कृत्वा सर्ववेदयज्ञक्रियाकरणकर्मारम्भाः शुभाशोभनाः प्रवर्तन्ते तमहमोङ्कारमादिं कृत्वा ऋग्यजुस्सामाशीर्वचनं बहुहृष्यमतं संविज्ञातं भवद्भिरनुज्ञातः पुण्यं पुण्याः कालान् वाचयिष्ये वाच्यताम्। ॐ भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवांसस्तनूभिर्व्यशेम देवहितं यदायुः। ॐ द्रविणोदा द्रविणसत्सुरस्य द्रविणोदासनरस्य प्रहिंसत द्रविणोदा वीरवती मिषन्नो द्रविणोदा रासते दीर्घमायुः। ॐ सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविताधरात्तात् सविता न स्वतु सर्वतातिं सविता नो रासतां दीर्घमायुः। ॐ नवो नवो भवति जायमानोऽह्नां केतुरुगतामेत्यग्रं भागं देवेभ्यो विदधात्यायन् प्रचन्द्रमातिरते दीर्घमायुः। ॐ उच्चादिविदक्षिणावन्तो सूर्ये अश्वदासह ते सूर्येण हिरण्यदामृतत्वं भजन्ते वासो दासोम प्रतिरन्त आयुः। ॐ आपमुन्दन्तु दिवसे दीर्घायुत्वाय वर्चसे यस्त्वा कीर्णामन्यमानः मर्त्यमर्त्योजोह विमे जातवेदो यशोऽस्मासु धेहि प्रजाभिरग्निमृतत्वमश्यां यस्मै त्वं सुकृते जातवेदौ लोकमग्ने कृणवस्योनम् अश्विनं सपुत्रिणं वीरवन्तं गोमन्तं रयिन्नाशतये स्वस्ति सन्त्वा सिञ्चामेजुषा प्रजामायुर्धनं च व्रत नियमतपस्वाध्याय क्रतुधमदानविशिष्टाः। तुम्ही लागी बशील बट ममा पाय पडा म्हणा भो ब्राह्मणाः मनः समाधीयतां समाहितमनसस्मः प्रसीदन्तु भवन्तः प्रसन्ना स्मः कलशोदकञ्चादाय तज्जलं यजमानहस्ते। यजमानीन पांच पांच एक चिपट 5 वेळ उदक घालचें यजमानाल हातार यजमानान तथास्तु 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 म्हणत उरचें। यजमान हस्ते शांतिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु शिवं कर्मास्तु कर्म समृद्धिरस्तु धर्म समृद्धिरस्तु वेद समृद्धिरस्तु शास्त्र समृद्धिरस्तु पुत्र समृद्धिरस्तु धन धान्य समृद्धिरस्तु इष्ट संपदस्तु बहिर्देशे सर्वारिष्ट निरसनमस्तु यत्पापं तत्प्रतिहतमस्तु यच्छ्रेयस्तरस्तु उत्तरे कर्मण्य विघ्नमस्तु उत्तरोत्तरमहरहरभिर्वृद्धिरस्तु उत्तरोत्तराः क्रियाः शुभाः शोभना सम्पद्यन्ताम् इष्टाः कामा सम्पद्यन्तां तिथिकरण मुहूर्त नक्षत्र संपदस्तु तिथिकरण मुहूर्त नक्षत्र ग्रह लग्नादिदेवता प्रियन्तां तिथिकरणे मुहूर्ते नक्षत्रे सगृहे सदैवते प्रियेतां दुर्गा पाञ्चाल्यो प्रियताम् अग्निपुरोगा विश्वे देवा प्रियन्ताम् इन्द्रपुरोगा मरुद्गणा प्रियन्तां ब्रह्मपुरोगा सर्वे वेदा प्रियन्तां विष्णुपुरोगा सर्वे देवा प्रियन्तां माहेश्वरी पुरोगा उमा मातरः प्रियन्तां वसिष्ठपुरोगा रहिणा प्रियन्ताम् अरुन्धती पुरोगा एकपत्न्य प्रियन्तां ऋषयः छन्दांसि आचार्या वेदा देवा यज्ञाश्च प्रियन्तां ब्रह्म च ब्राह्मणा च प्रियन्तां श्री सरस्वत्यो प्रियेतां श्रद्धा मेधे प्रियतां भगवती कात्यायिनी प्रियतां भगवती माहेश्वरी प्रियतां भगवती पुष्टिक्री प्रियतां भगवती तुष्टिक्री प्रियतां भगवती ऋद्धिक्री प्रियतां भगवती वृद्धिक्री प्रियतां भगवन्तौ विघ्नविनायकौ प्रियेतां भगवान् स्वामी महासेनः सपत्नीकः ससुतः सपार्षदः सर्वस्थानगतः प्रियन्तां हरिहर हिरण्यगर्भा प्रियन्तां सर्वा ग्रामदेवता प्रियन्तां सर्वा कुलदेवता प्रियन्तां सर्वा वास्तुदेवता प्रियन्तां बहिरपः हताः ब्रह्मद्विषः हताः परिपन्थिनः हताः अस्य क्रमणो विघ्नकर्तारः शत्रवः पराभवं शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वीतयः शुभानि वर्धन्तां शिवा आपः सन्तु शिवा ऋतवः सन्तु शिवा अग्नयः सन्तु शिवा आहुतयः सन्तु शिवा ओषधयः सन्तु शिवा वनस्पतयः सन्तु शिवा अतिथयः सन्तु अहोरात्रे शिवे स्यातां निकामे निकामेन पर्जन्यो वर्षतो फलिन्यो न ओषधयः पच्यन्तां योगक्षेमो नः कल्पतां शुक्राङ्गारकबुध बृहस्पति शनैश्चर राहु केतु सोम सहित आदित्य पुरोगाः सर्वे ग्रहाः प्रीयन्तां भगवान् नारायण प्रीयतां भगवान् पर्जन्यः प्रीयतां प्रीयतां भगवान् स्वामी महासेनः पुण्यं पुण्याहं वाचयिष्ये। वाच्यताम्। ओम उद्गातेव शकुने सामगायसि ब्रह्मपुत्रे वसवने शुशंससि वृषेव वादे शिशुमतिरपीत्या सर्वतो नः शकुने भद्रमावद विश्वतो नः शकुने पुण्यमावद याज्यया यति पितृवै याज्या पुण्यैव लक्ष्मीं पुण्यामेव तल्लक्ष्मीं संभावयति पुण्यां लक्ष्मीं संस्कुरुते। ओम यत्पुण्यं नक्षत्रं तद्वत्कुर्वीतोपव्यूषं यदा वै सूर्य उदयति अथ नक्षत्रं नेति यावति तत्र सूर्यो गच्छेत यत्र जघन्यं पश्येत तावति कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते। तानि वा एतानि यमनक्षत्राणि यान्येव देवनक्षत्राणि तेषु कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते। मह्यं मणा सहकुटुम्बिने महाजनान् नमस्कुर्वाणाय आशीर्वचनोपेक्षमाणाय अद्य करिष्यमाण संकल्पित लघुविष्णु जप होम विधानांग संकल्पित कर्मणः पुण्याहं भवन्तो ब्रुवन्तु। अस्तु पुण्याहं पुण्याहं भवन्तो ब्रुवन्तु। ओम पुण्याहं भवन्तो ब्रुवन्तु। ओम स्वस्तये वायुमुपब्रवामहै सोम स्वस्ति भुवनस्य स्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः। आदित्य उदयनीयः पथ्ये वेतः स्वस्त्या प्रयन्ति पथ्यां स्वस्तिमभ्युद्यन्ति स्वस्त्ये वेतः प्रयन्ति स्वस्त्युद्यन्ति स्वस्त्युद्यन्ति। ओम स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु। ओम अष्टौ देवा वसवः सौम्यासः चतस्रो देवीररात्रविष्टाः ते यज्ञं पान्तुरजसः परस्तात् संवत्सरिणमृतग स्वस्ति मह्यं सहकुटुम्बिने महाजनान् नमस्कुर्वाणाय आशीर्वचनोपेक्षमाणाय अद्य करिष्यमाण संकल्पित लघुविष्णु जप होम विधानांग संकल्पित कर्मणः कर्मणि ओम स्वस्ति भवन्तो ब्रुवन्तु। ओम स्वस्ति भवन्तो ब्रुवन्तु। ओम स्वस्ति भवन्तो ब्रुवन्तु। ओम ऋद्ध्यामस्तोमं सनुयाम वाजमानो मन्त्रं सरथेहोपयातं यशो न पक्वं मधुगोष्वन्तरा भूतांशो अश्विनो काममुप्राह सर्वां वृद्धिमृद्ध्यामिति तं वै तेजसैव पुरस्तात्पर्यभवच्छन्दोभिर्मध्यतो अक्षरैरुपरिष्टात् गायत्र्या सर्वतोद्वारचाहं परिभूय सर्वां वृद्धिमार्ध्नोत् सर्वां वृद्धिमृध्नोति य एवं वेद। ओम वृद्ध्यास्म हव्ये नमसोपसद्या मित्रं देवं मित्रधेयन्नो अस्तु अनुराधानभिषा वर्धयन्तः शतं जीवेम शरदः सवीराः। त्रीणि त्रीणि वै देवानां वृद्धानि त्रीणि छन्दागोसि त्रीणि सवनानि त्रय इमे लोकाः ए वृद्ध्यामेव तद्वीर्य एषु लोकेषु प्रतितिष्ठति। मह्यं सहकुटुम्बिने महाजनान् नमस्कुर्वाणाय आशीर्वचनोपेक्षमाणाय अद्य करिष्यमाण संकल्पित महाविष्णु जप होम विधान मध्ये प्रत्येकं लघुविष्णु विधानांग संकल्पोक्ताख्यस्य कर्मणः ऋद्धिं भवन्तो ब्रुवन्तु। ऋद्धिं भवन्तो ब्रुवन्तु। ओम ऋद्धिं भवन्तो ब्रुवन्तो। दिवलेक हळदी कुमकुम लाया यजमानी। ओम यजमाना नक्षत्र घालचे दिवलेचेर। ओम श्री जात श्रिय आनिर्याय श्रियं वयोचरितृभ्यो ददाति श्रियं वसानामृतत्वमायन भवन्ति सत्या समिधामितद्रौ श्रिय एवैनं तच्छ्रियामा ददाति सन्ततमृचावषट्कृत्यं सन्तत्यै सन्धीयते प्रजया पशुभिर्य एवं वेद। ओम यस्मिन् ब्रह्माभ्यज यत्सर्वमेतत् अमुञ्च लोकमिदमुच्च सर्वं तन्नो नक्षत्रमभिजिद्विदित्या श्रन्द्रहातृणीयमानम् अहेबुज्ञमन्त्रं मे गोपाय मृगयत्र विदाविदुः ऋचः सामान्यजुह्वी साहि श्रीरमृता सतां मह्यं मणा सहकुटुम्बिने महाजनान् नमस्कुर्वाणाय आशीर्वचनोपेक्षमाणाय अद्य करिष्यमाण महाविष्णु जप होम विधानांग प्रत्येकं संकल्पित लघुविष्णु जप होम विधानांग संकल्पोक्ताख्यस्य कर्मणः श्रीः अस्तु इति भवन्तो ब्रुवन्तु। श्रीरस्त्विति भवन्तो ब्रुवन्तु। श्रीरस्त्विति भवन्तो ब्रुवन्तु। यजमानस्य गोत्राभिवृद्धिरस्तु कर्माङ्गदेवता श्रीलक्ष्मीनारायणः प्रीयताम्। ओम शुक्रेभिरङ्गैरज आततन्वान् कृतुं पुनः कविभिः पवित्रैः शोचिर्वसानः पर्यायुरपां श्री ओमिमे ते बृहतीरनूनाः तदप्येकत्लोको भगीतो मरुतः परिवेष्टारो मरुत्तस्यावसङ्ग्रहे आविक्षितस्य कामप्रेर्विश्वे देवा सभासद इति उत्तरकलशं दक्षिणहस्ते दक्षिणकलशं वामहस्ते गृहीत्वा ताभ्यां धाराद्वयं सन्ततं पात्रे निषिञ्चेदेभिर्मन्त्रैः ओम वास्तो पते प्रतिजानि हस्मान् त्वा वेचो अनमिवो भवानः यत्त्वेम हे प्रतिधन्नो जुषस्वजन्नो भवद्विपदे खञ्चरुपदे वास्तोपदे प्रतरणो नेधिगयस्पानो गोभिरश्वेभिरिन्दो अजरा स्वस्ते सख्ये श्यामपि देव पुत्रान् प्रतिनो जुषस्व वास्तोपदे शग्मया संसदाचे सखीमहिरणमया गातुमत्या पाहि क्षेमहुतयोगे वरुन्नो यूयं पात स्वस्तिभिः सदा नः। ओममेव वास्तोपदे विश्वारूपाण्या विशन्न सखा सुचेव येधिनः मणा शिवं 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 कर्तुर्वामतः पत्नीमुपवेश्य। ओम बायल एक दाव्यान घेऊन बसा. होमकुंडाक तुमगेले यज्ञाच परिसरांत उदा प्रोक्षण करून घ्या. ओम समुद्रज्येष्ठा सलिलस्य मध्यात् पुनानायन्त्यनिविशमानाः इन्द्रो या वज्रीवृषभोररारुता आपो देवीर्हमा भवन्तो. ओम या आपो दिव्यावत वा स्रवन्ति खनित्रीमावत वा या स्वयञ्जाः समुद्रार्थाया शुचयः पावकास्ता आपो देवीर्हमा भवन्तो. यासां राजा वरुणो याति मध्ये सत्यान्द्रते अवपश्यञ्जनानां मधुश्च्युत शुचयो या पावकास्ता आपो देवीर्हमा भवन्तो. यासु राजा वरुणो यासु सोमो विश्वे देवाया सूर्यं वदन्ति वैश्वानरो या स्वग्निप्रविष्टतापो देवीर्हमामवन्तो. त्रायन्तामिह देवा त्रायतामृताङ्गणः त्रायन्तां विश्वा भूतानि यथायमरपासत आपहिद्वा उभे खजीरापो चातनेः आप सर्वस्य भेषजेस्तास्ते कृण्वन्तु भेषजं हस्ताभ्यां दश शाखाभ्यां जिह्वा वाचः पुरोगवे अनामयत्नोभ्यां त्वा ताभ्यान्तोपस्पृशामते. इमा आपश्यवतमा इमा सर्वस्य भेषजीः इमा राष्ट्रस्य वर्धनिरिमा रात्रभृतोऽमृताः याभिरिन्द्रमभ्यषिञ्चत् प्रजापति सोमं राजानं वरुणयमं मनुं ताभिरद्भिरभिषिञ्चामि त्वामहं राज्ञां त्वमधिराजो भवेह महान्तं त्वामहीनां सम्राजं चर्हिणीनां देवी जनित्रेजि जनत भद्रा जनित्रेजि जनत. ओम देवस्य त्वा सवितुः प्रसवेश्वनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् अग्नेस्तेजसा सूर्यस्य वर्चसेन्द्रस्येन्द्रियेणाभिषिञ्चामि बलाय श्रिययेषसेन्नाद्याय. ओम भूर्भुवस्वरमृताभिषेकोऽस्तु शान्तिः पुष्टिस्तुष्टिश्चास्तु तथास्तु. म्हणा पवित्र काढा. पहिले वारी बसा, पहिले वारी बसा. पवित्र होय. यत्वगस्थिगतं पापं देहे तिष्ठति मामके प्राशनात् पञ्चगव्यस्य दहत्यग्निर्वेन्धनं प्रथमं पञ्चगव्यं तदनन्तरं तीर्थम्. प्रथमं कायशुद्ध्यर्थं द्वितीयं धर्मसाधनं तृतीयं मोक्षदं प्रोक्तं विप्रमन्त्रोदकं शुभम्. ओम आमूरजः प्रत्यावर्तयेमा केतुमद्दुन्दुभिर्वावदीति समश्वपर्णाश्चरन्ति नो नरोत्माकमिन्द्ररथिनो जयन्तु. मणा पुण्याः वाचन फल समृद्धिः अस्तु इति भवन्तो ब्रुवन्तु. पुण्याः वाचन फल समृद्धिरस्तु. पवित्र घालून घेतलं नाही. आचा होय हात धुवून घ्या, पवित्र घालून घ्या. आचार्यादिरत्वे वर्णन करिष्ये. यजमानाला गोत्र उच्चार करा. मया म्हणा मया संकल्पित लघुविष्णु जपहोम विधान कर्मणि यथोक्त कर्म कर्तुम. भटमाल गोत्र तुम्हाला म्हणा आचार्यं त्वाम अहं व्रणे. दोन्ही हातान देऊ का? दोन्ही हातान. व्रतोऽस्मि यथा ज्ञानतः कर्म करिष्यामः. नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाशिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः. भटमामा पाय पडा बशीलकडे नाही. म्हणा अस्य यागस्य निष्पत्तौ भवन्तः अभ्यर्थिताः मया सुप्रसन्नाः प्रकुर्वन्तु कर्मेदं विधिपूर्वकं. सर्व ब्राह्मणाला विनंती करून घ्या बरे रीतीने हे कार्य करून देऊ का म्हणून. भटमाम सांगताचे सर्व तुमगे लागेल लागेल पुरा भटमामाला अभिप्राय हा व्यक्ला सांगतात. कुठलो काल मनात तेंचे सा हां. यथाज्ञानतः कर्म करिष्यामः. जे एक यज्ञाराधना पूजा अर्चन हे कशी कर का म्हणले बदल आमकां गुरु मठान तो उपदेश जाल्लो आसा मंत्रोपदेश. ते खंयचे कर्मांग हे आयचे दिवसा तुमी लघु विष्णु विधान दवरलें आसा. हे आमी सीतापती रामचंद्राले वीरविठ्ठलाले की सर्व मेळून आमी प्रार्थना केल्या वय नवें देवाले प्रार्थना केलें यजमानाले सर्व. अभीष्ट सिद्धी जावका, सर्व अरिष्ट निवारण जावका, सर्व पाप परिहार जावका। तुवें आमकां वैदिकांक यजमानांक बुद्धी प्रेरणा दिवन तूं संप्रीत जाव तशें हें कार्य करून घेवका म्हूण आमी देवाले प्रार्थना केल्या वीरविठ्ठलाले। म्हण आपणें आमी ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं म्हूण सांगता कृष्ण परमात्मो। जे आपणेचेर विश्वासू, आपणेचेर श्रद्धा, आत्म्याचेर एक आत्मीयता दवरता तेच प्रमाणारे आपूण आपणाले भजकाले भक्ताले सर्व अभीष्ट सिद्धी करता अशें म्हूण सांगलें। तेच प्रमाणार तुमी स्वाम्याल उपस्थिती आनी हो एक श्रावण मासांतलो पर्व कालो आनीक विशेष जावन विष्णू उपासनेक योग्य जावन आशिल्लो हो म्हयनो मास आनीक तस्सल एक दिवसा भितर तुमी आजी वेंकटरमणाल दिवस शनिवार स्थिरवार तस्सल दिवसान तुमकां योगायोगान प्रत्येकल्यान तुमकां एक लघु विष्णु विधान करता तसले एक अवकाशो तुमी केल्ले संपादन केल्ले धनांचो विनियोग करचे हो एक पुण्यतम पर्वकाल तुमकां दिल्लो आसा। आमी देवाले प्रार्थना केल्या तेच प्रमाणान आमकां आमी नमगल देव आमकां तुमगेले यजमानान बरेपण कोरगेन बरेपण जावचें तशी हें कार्य कशी कर का म्हणून देवा आमी सांगलें की तो देव आमकां प्रेरण दितलोचे। हें सर्व तुमगेलें कर्तव्य यज्ञाराधना दिल्ली जबाबदार आमी देवाचेर दवरल्या। देव आमकां प्रेरणा सूचना दिल्ले प्रमाणे हें कार्य करून तुमी आमकां आतां सुपार दिल्या न्ही, हीची सुपार आमी तुमकां कडेर दिवची। देवाले प्रार्थना करून प्रसाद दिताचे तशी तो तांस्तथैव भजाम्यहं तुमगेलें कार्य तुमगेलो संकल्प तुमगेले मनांतली इच्छा कसल आसा ती सर्वसिद्धी जाव तशी देव अनुग्रह करो म्हणून सर्व ब्राह्मण बरे रीतीन करून दिता म्हणून तुमकां आश्वासन दिता। यांतु देवगणा सर्वे पूजामादाय पार्थिवीम् इष्टकाम प्रसिद्ध्यर्थं पुनरागमनाय च आवाहित महागणपतिं वरुणं च विसर्जयामि। यजमानान थंय बसून गायत्री जप की करच्यो। बायलांनी श्रीराम जय राम जय जय राम कोणे उल्लोच ना, श्री नामस्मरण करा। वैदिकान कोणे कर्मांक करता आशिल्लें आतां हे न्यास संकल्प ध्यान करून न्हू सुरू करका। सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो गुरुभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। ओम श्री केशवाय नमः, ओम नारायणाय नमः, ओम माधवाय नमः, ओम गोविंदाय नमः, ओम विष्णवे नमः, ओम मधुसूदनाय नमः, ओम त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षजाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्री कृष्णाय नमः। पुनराचम्य ओम श्री केशवाय नमः, ओम नारायणाय नमः, ओम माधवाय नमः, ओम गोविंदाय नमः, ओम विष्णवे नमः, ओम मधुसूदनाय नमः, ओम त्रिविक्रमाय नमः, ओम वामनाय नमः, ओम श्रीधराय नमः, ओम ऋषिकेशाय नमः, ओम पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षजाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः। पवित्रं धृत्वा प्रणवस्य परमेष्ठि परब्रह्मर्षि परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः। ओम भूः ओम भुवः ओम स्वाहा ओम महः ओम जनः ओम तपः ओम सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। आपो ज्योतिरसमृतं ब्रह्म भूर्भुवस्वरों वर्तमाने भक्तु नाम संवत्सरे दक्षिणायने वर्षऋतौ अधिन्दिज श्रावणमासे शुक्लपक्षे अद्य चतुर्थ्याम् अद्य वासनः स्थिरवासरयुक्तायां विष्णुनक्षत्रे विष्णुयोगे विष्णुकर्णे एवं गुणविशेषेण विशिष्टायां शुभपुण्यतिथौ श्रीमन्मध्वाचार्याणां हृत्कमलमध्ये निवासे अनन्तकल्याण गुणपरिपूर्ण क्षीराधीशायी श्रीमद्वल्लभ श्री विष्णुप्रेरण्या ऋणप्रीत्यर्थं मया मणा संकल्पित यजमानेन संकल्पित लघु विष्णुविधान कर्मणे व्रतोऽहं आचार्योचित कर्म करिष्ये तदंग अधिकार सिद्ध्यर्थं भूतोच्चाटन आसन दिग्बंधन गुरु नमस्कार दाहन करिष्ये पूजाधिकार्थं करिष्ये तदंग पंचामृतानि पूजानि च करिष्ये। अतः अपसर्पमधिभूतोजाटनमन्त्रस्य मम शरीरस्य शिरसि स्मृतिश्छन्दः मुखे सद्यो देवतारदये समस्तभूतोजाटनयोगः। ओम अपसर्पमये भूताये भूताभूताः ये भूताभूतानस्ते गच्छन्ति अपक्रामन्तु भूतानि भूताच्युताः तेषामभ्यारोधेन यज्ञकर्मस्मारभे छोटियामुद्रया वामभागे सहाये सर्वजाटनमन्त्रात्मा आसनं परिकल्पनं पृथ्वी पृथ्वी मेरु शिरसि कूर्मो देवतारदये छन्दः मुखे आसे योगः। ओम पंचधारयमारयमारयमावित्रं गुरुजासनं आसनं माञ्जभूतभूधरे दुधरे दुधां सुरें श्री ओम निरस्तनिरावसुः वपुपप्रच्य इदमाश्रये सनासनासीदामि आसने आसने धरे स्कन्धे स्कन्धे मे इत्यासनं आसनं ओम भूः इत्यासनं ओम भूः स्वरोम इत्यासनं ओम मम मम नमः नमः कूर्माय नमः वराहाय नमः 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 कामकाराय नमः ओम मम वज्राय नमः नमः ओम अस्त्राय फट फट इति नारायणाय ब्रह्मणं कृत्वा ओम ब्रह्मोरारावचिरान्धये नमः राकारावचिरान्धिन्यात्वा ओम ऐन्द्यानि बध्नामि ओम नमश्चन्द्राय स्वाहा चक्रनिजां प्रदर्श्य सर्वादिशो वदिशोयात् ओम गुरुं पूर्वं गुरुं मध्यं व्यासं व्याधिं सरस्वतीं बाणाजोषी हरिं हेमन्द्रेशं वासुदेवकं श्री गुरुभ्यो नमः परमगुरुभ्यो नमः श्रीमद्तीर्थ भगवत्पादाचार्य गुरुभ्यो नमः ओम वेदव्यासाय नमः भारत्याय नमः सरस्वत्यै नमः ओम वायवे नमः ओम ब्रह्मणे नमः। ओम यम ओम इति षड्वा षड्वा ओम यम ओम ओम यम ओम यम ओम यम ओम यम ओम ओम यम ओम तं शुष्कं भावयेत हृदयमानय हृदये त्रिकोणमण्डलमध्यस्थः रक्तवर्णः अग्न्यायामि श्री संकीर्णो भगवान् मच्छरीरस्थं पुरुषं अग्निनादिनहतो ओम रम ओम इति द्वादशवार ओम रम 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 तद्भस्मवामनासानासेन बहिर्निस्सारयेत शिरसि शिरसि मण्डलमध्यस्थः वेदं वेदं यामि यामि श्री वासुदेवो भगवान् अमृतवृष्ट्या वरुणेन ओम ओम इति चतुर्विंशतिवार ओम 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 ब्रह्म ब्रह्म ओम नारायणाय ओम मूलेन प्राणायामः ओम ओम भूम हृदयाय नमः ओम। स्वाहा स्वाहा ओम स्वाहा सूर्यात्मने संकर्षणाय शिखायोषड ओम भूर्भुव स्वाहा प्रजापत्यात्मने श्रीवासुदेवाय कवचाय हुम सत्यं नारायणाय अस्त्राय फट एतेषां तत्त्वमन्त्राणाम् अन्तर्यामि ऋषि शिरसे दैवी गायत्री छन्दामुखे श्रीलक्ष्मण श्रीशक्त्यादि तत्त्वरूपी श्रीलक्ष्मीनारायणो देवता हृदये मात्रका तत्त्वन्यासे विनियोगः प्रधानोपमवर्णानि द्विभुजान्यप्यशेषतः कृताञ्जलिपुटानेव प्रधानन्तं हरिं प्रति ओम पराशक्त्यादि तत्त्वरूपी श्रीलक्ष्मीनारायण प्रेरणया तत्त्वादि तत्त्वन्यासे विनियोगः ओम पराय शक्त्यात्मने श्रीलक्ष्मीनारायणाभ्यां नमः ओम पराय प्रतिष्ठात्मने श्रीलक्ष्मीनारायणाभ्यां नमः ओम पराय संविदात्मने श्रीलक्ष्मीनारायणाभ्यां नमः ओम पराय स्फूर्त्यात्मने श्रीलक्ष्मीनारायणाभ्यां नमः ओम पराय प्रवृत्त्यात्मने श्रीलक्ष्मीनारायणाभ्यां नमः ओम पराय विद्यात्मने श्रीलक्ष्मीकलात्मने विद्यात्मने श्रीलक्ष्मीनारायणाभ्यां नमः ओम पराय मत्यात्मने श्रीलक्ष्मीनारायणाभ्यां नमः ओम पराय नियत्यात्मने श्रीलक्ष्मीनारायणाभ्यां नमः ओम पराय मायात्मने श्रीलक्ष्मीनारायणाभ्यां नमः ओम पराय पुरुषात्मने ब्रह्मवायुभ्यां नमः ओम पराय अव्यक्त्यात्मने ब्रह्माणि भारतीभ्यां नमः ओम पराय महदात्मने ब्रह्मवायुभ्यां नमः वाम वाम बाहौ ओम पराय अहंकारात्मने गरुडशेषरुद्रेभ्यो नमः दक्षिणोरौ ओम पराय मन आत्मने स्कन्देन्द्राभ्यां नमः वामोरौ ततो दक्षिणहस्ताङ्गुष्ठादिपञ्चाङ्गुलीषु ओम पराय श्रोत्रात्मने दिग्देवताभ्यो नमः ओम पराय त्वगात्मने प्राणाय नमः ओम पराय चक्षुरात्मने सूर्याय नमः ओम पराय जिह्वात्मने वरुणाय नमः ओम पराय घ्राणात्मने अश्विभ्यां नमः ततो वामहस्ताङ्गुष्ठादिपञ्चाङ्गुलीषु ओम पराय वागात्मने वह्नये नमः ओम पराय पाण्यात्मने दक्षाय नमः ओम पराय पादात्मने जयन्ताय नमः ओम पराय पायवात्मने मित्राय नमः ओम पराय उपस्थात्मने मनवे नमः ततो दक्षिणपादाङ्गुष्ठादिपञ्चाङ्गुलीषु ओम पराय शब्दात्मने बृहस्पतिप्राणाभ्यां नमः ओम पराय स्पर्शात्मने अपानाय नमः ओम पराय रूपात्मने व्यानाय नमः ओम पराय रसात्मने उदानाय नमः ओम पराय गन्धात्मने समानाय नमः ततो वामपादाङ्गुष्ठादिपञ्चाङ्गुलीषु ओम पराय आकाशात्मने महागणपतये नमः ओम पराय वायवात्मने वायवे नमः ओम पराय तेजात्मने वह्नये नमः ओम पराय अभात्मने वरुणाय नमः ओम पराय पृथिव्यात्मने शनैश्चरद्राभ्यां नमः ओम ओम नमो नारायणाय ओम ओम भूः अग्न्यात्मने अनिरुद्धाय नमः अनिरुद्धाय हृदयाय नमः ओम भुवः वायुवात्मने प्रद्युम्नाय हृदये स्वाहा ओम स्वाहा सूर्यात्मने संकर्षणाय शिखाय उघड ओम भूर्भुवः स्वाहा प्रजापत्यात्मने वासुदेवाय कवचाय हुम ओम सत्यं नारायणाय अस्त्राय फट ओम एतेषां मातृकामन्त्राणाम् अन्तर्यामि ऋषि शिरसि दैवी गायत्री छन्दः मुखे श्री अजादिरूपी श्री लक्ष्मीनारायणो देवता हृदये मातृकान्यासे विनियोगः ओम उद्यद्भास्वसमाभा सच्चिदानन्देकदेहवान् चक्रशङ्खगदा पद्मधरोध्येयोऽहमीश्वरः लक्ष्मीधराभ्यां माश्लिष्टस्वमूर्तिगणमध्यगः ब्रह्मवायुशिवाईश विपैशक्राधिकैरपि सेव्यमानोऽधिकं भक्त्या नित्यनिःशेषशक्तिमान् मूर्तविष्टापि ध्येयाश्चक्रशङ्खवराभयैः युक्ताः प्रदीपवर्णाश्च सर्वाभरणभूषिताः तादृग्रूपा च पञ्चाशत् ज्ञानमुद्रा भयोदिताः तङ्कीदण्डी च धन्वी च तत्तद्युक्ता स्वामतः ध्याये नृसिंहं रुवृत्रवित्नेतं जानुप्रसक्तकरयुग्ममथापराभ्यां चक्रन्दरं च दधतं प्रियया समेतं दिग्मांशुकोट्यधिकतेजसमग्र्यशक्तिम् अजादिरूपी श्रीलक्ष्मीनारायण प्रेरणया अजादिरूपी लक्ष्मीनारायण प्रीत्यर्थं मातृकान्यासं करिष्ये। ओम ओम अम्मजाय नमः शिरसि ओम आमानन्दाय नमः सर्वस्मिन् मुखे ओम इं इन्द्राय नमः दक्षिणनेत्रे ओम ईं ईशाय नमः वामनेत्रे ओम उं उग्राय नमः दक्षिणकर्णे ओम ऊं ऊर्जाय नमः वामकर्णे ओम ऋं ऋतुम्भराय नमः दक्षिणनासापुटे ओम ऋं मृगाय नमः वामनासापुटे ओम नृं नृषाय नमः दक्षिणकोले ओम नृं नृजये नमः वामकपोले ओम एं एकात्मने नमः ऊर्ध्वोष्ठे ओम ऐं ऐराय नमः अधरोष्ठे ओम ॐ ओजोवृते नमः ऊर्ध्वदन्तपङ्क्तौ ओम औं औरसाय नमः अधोदन्तपङ्क्तौ ओम अं अन्ताय नमः मूर्ध्ने ओम अह अर्धगर्भाय नमः वाचि ततो दक्षिणबाहु सन्धिचतुष्टये अग्रे च ओम कंकपिलाय नमः ओम कंखपतये नमः ओम गंगरुडासनाय नमः ओम घंघर्माय नमः ओम गंगसाराय नमः ततः वामबाहु सन्धिचतुष्टये अग्रे च ओम चञ्चार्वङ्गाय नमः ओम छं छन्दोगम्याय नमः ओम जञ्जनार्दनाय नमः ओम झञ्झाडितारे नमः ओम ञञ्यमाय नमः ततो दक्षिणपाद सन्धिष्वग्रे च ओम टण्टङ्किने नमः ओम ठण्ठलकाय नमः ओम दण्डरकाय नमः ओम ढण्ढरिणे नमः ओम नन्नात्मने नमः। ततो वामपादसन्धिष्वग्रे च ॐ तन्ताराय नमः ॐ थन्थपाय नमः ॐ दण्डिने नमः ॐ धन्धन्मिने नमः ॐ नन्दम्याय नमः ॐ पम्पराय नमः दक्षिणकुक्षौ ॐ फं फलिने नमः वामकुक्षौ ॐ बम्बलिने नमः पृष्ठे ॐ भं भगाय नमः गुह्ये ॐ मम्मनवे नमः तुन्दे ॐ यं यज्ञाय नमः हृदये ॐ रं रामाय नमः त्वचि ॐ लं लक्ष्मीपतये नमः चर्मणि ॐ वंवराय नमः मांसे ॐ शं शान्तसंविदे नमः रुधिरे ॐ शं षड्गुणाय नमः मेधसे ॐ संसारात्मने नमः मज्जायाम् ॐ हं हंसाय नमः अस्ति सन्दिशो ॐ लं लालुकाय नमः प्राणे ॐ क्षं नृसिंहाय नमः जीवे। अनेन मातृकान्यासेन श्रीलक्ष्मीनारायणप्रियतां कृष्णार्पणमस्तु। ॐ ॐ नमो नारायणाय ॐ मूलेन प्राणायामः ॐ ॐ क्रुद्धोलकाय हृदयाय नमः ॐ महोलकाय तर्जनीभ्यां श्रुते स्वाहा ॐ वीरोलकाय मध्यमाभ्यां शिखावुषड ॐ द्युल्काय अनामिका बहुकचायुं सहस्रोलकाय करतलकर्विष्टाभ्यां अस्त्राय फट ॐ ॐ विश्वाय नमः शिरसे ॐ नन्तैजसाय नमः नेत्रयोः ॐ प्राज्ञाय नमः नासायां नान्तुर्याय नमः वाचि ॐ राम आत्मने नमः हृदि ॐ यम् अन्तरात्मने नमः नाभौ नाम परमात्मने नमः जान्वोः यं ज्ञानात्मने नमः पादयोः। ॐ यस्य श्रीनारायणाष्टाकरमन्त्रस्य अन्तर्यामि ऋषि शिरसि दैवी गायत्री छन्दः मुखे श्रीलक्ष्मीनारायणो देवता हृदये यथाशक्तिमूलमन्त्रजपे विनियोगः। ॐ उद्यद्भात्वसमाभासच्चिदानन्देकदेहवान् चक्रशङ्खगदा पद्मधरोध्येयोऽहमीश्वरः लक्ष्मीधराभ्यां मातृष्टत्वमूर्तिगणमध्यगः ब्रह्मवायुशिवायिश विपैशक्रादिकैरपि सेव्यमानोऽधिकं भक्त्या नित्यनिःशेष शक्तिमान् मूर्तयोष्टापि ध्येयाश्चक्रशङ्खवराभयैः युक्ताः प्रदीपवर्णाश्च सर्वाभरणभूषिताः पूजाधिकारसिद्ध्यर्थम् 28 वारं मूलमन्त्रजपाख्यं कर्म करिष्ये। ॐ ॐ नमो नारायणाय ॐ ॐ क्रुद्धोलकाय हृदयाय नमः महोलकाय हृदये स्वाहा वीरोलकाय शिखावृष्टद्युल्काय कवचाय हुं सहस्रोलकाय त्राय फट ॐ ॐ विश्वाय नमः शिरसि नन्तैसान् नेत्रयोः ॐ प्राज्ञाय नमः नासायां नान्तुर्याय नमः वाचि राम आत्मने नमः हृदयं मन्त्रात्मने नाभौ नाम परमात्मने जान्मोः। अस्य श्रीनारायणाष्टाकरमन्त्रस्य अन्तर्यामि ऋषि शिरसि दैवी गायत्री छन्दः मुखे सवित्रनामक श्रीलक्ष्मीनारायणो देवता हृदये ॐ उद्यद्भाससमाभासच्चिदानन्देकदेहवान् चक्रशङ्खगदा पद्मधरोध्येयोऽहमीश्वरः लक्ष्मीधराभ्यां मातृष्टस्वमूर्तिगणमध्यगः ब्रह्मवायुशिवायीश विपैशक्रादिकैरपि सेव्यमानोऽधिकं भक्त्या नित्यनिःशेषशक्तिमान् मूर्तयोष्टापि ध्येयाश्चक्रशङ्खवराभयैः युक्ताः प्रदीपवर्णाश्च सर्वाभरणभूषिताः। अनेन यथाशक्तिपूजाधिकारसिद्ध्यर्थं यथाशक्तिमूलमन्त्रजपाराधनेन भगवान् सवित्रनामक श्रीलक्ष्मीनारायणप्रिय श्री मुख्यप्राणान्तर्गतलक्ष्मीनारायणप्रियतां तत्सत् श्री कृष्णार्पणमस्तु। ॐ स्वस्यय अनन्तार्क्ष्यमरिष्टनेमिं महद्भूतं वायसं देवतानाम् असुरघ्नमिन्द्रसुखं समत्सु बृहद्यशो नावमिवारुहेमा औं होमुच माङ्गिरसङ्गयं च स्वस्यात्रेयं मनसा च तार्क्ष्यं प्रयतपाणिशरणं प्रपद्ये स्वस्य सम्बाधे शुभयन्वस्तु। देवाः अयान्तु यातु धानापयान्तु विष्णोर्देवयजनं रक्षस्व भूमो प्रादेशं कुर्यात्। कलशजले गन्धपत्र तुलसीदलं निधाय हस्तन्निधाय ॐ कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणासुताः कुक्षौ च सागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो हेतर्मणः अङ्गैश्च सहिता सर्वे कलशां वसुमाश्रिताः। अत्र गायत्री सावित्री शान्तिः पुष्टिकरी तथा आयान्तु देव पूजार्थं दुरितक्षयकारकाः सर्वे समुद्राश्रितस्तीर्थानि जलदानदाः आयान्तु देव पूजार्थम् अभिषेकार्थसिद्धये। ॐ इमं मे गङ्गे यमुने सरस्वती शुतोदृस्तोमं स च तापरुष्णिया असिक्नियाम रुद्रदेवतस्य यार्जिकी ये शृणुया व्योमया सीता सीते सरित यत्र सङ्गथे तत्राप्लुतासो दिवमुत्पतन्ति एवैतन्वां विसृजन्ति धीरास्ते जनासोऽमृतत्वं भजन्ते या प्रवतो निवत उद्वत उध्वन्वतीर्णुदकाश्चयाः ता अस्मभ्यं वयसापि नवमाना शिवा देवीर शिपदा भवन्तु सर्वा नद्यो विश्विदा भवन्तु। कलशदेवताभ्यो नमः। निर्विषीकरणार्थं तार्क्ष्यमुद्रा अमृतीकरणार्थं धेनुमुद्रा पवित्रीकरणार्थं शङ्खमुद्रा दिग्बन्धनार्थं गदामुद्रा। महामुद्रां संरक्षणार्थं चन्द्रमुद्रां चक्रमुद्रामिति पञ्चमुद्रा प्रदर्श्य अष्टवारं मूलेनाभिमन्त्र्य। ॐ कलशकीर्तिमायुष्यं प्रज्ञां मेधां श्रियं बलं योग्यतां पापहानिं च पुण्यवृद्धिं च साधयेत। सर्वक्षेत्रमयो यस्मात् सर्वतीर्थमयो यतः अतो हरिप्रियोऽसि त्वं पूर्णकुम्भ नमोऽस्तु ते। कलशदेवताभ्यो नमः। प्रार्थनां समर्पयामि। अनेन कलशपूजाराधनेन भगवान् तेन श्रीलक्ष्मीनारायणप्रियतां कृष्णार्पणमस्तु। ॐ शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवतं पृष्ठे प्रजापतिं विन्द्यादग्रे गङ्गा सरस्वती त्रिलोक्यां यानि तीर्थानि वासुदेवत्न्यसाज्ञया शङ्खे तिष्ठन्ति विप्रेन्द्रं तस्मात् शङ्खं प्रभूजयेत। ॐ त्वं पुरा सागरोत्पन्नो विष्णुना विधृतकरे नमितः सर्वदेवैश्च पाञ्चजन्य नमोऽस्तु ते। दर्शनेन शङ्खस्य किं पुनः स्पर्शने युतो विलयं यान्ति पापानि सिंहवद्भास्करोधये। ॐ पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्खः प्रचोदयात्। ॐ पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्खः प्रचोदयात्। ॐ पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नः शङ्खः प्रचोदयात्। ॐ शङ्ख पद्म गरुड सुरभिमुद्रा प्रदर्श्य अष्टवारं मूलेनाभिमन्त्र्य शङ्खदेवताभ्यो नमः। सकलपूजार्थे गन्धाकदपुष्पं समर्पयामि। शङ्खजलेन अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरशुचिः। ॐ मध्ये क्षीरं दुदध्यादिन्यसेत् पूर्वादिकुमात् दधिवामनदैवत्यं गोविन्दं क्षीरमेव च आद्यं च विष्णुदैवत्यं मधुनि मधुसूदनं शर्करा चाच्युतं विन्द्यादेताः पञ्चामृतदेवताः। पञ्चामृतदेवताभ्यो नमः। सर्वोपचारार्थे गन्धाखदपुष्पं समर्पयामि। ॐ अथ घण्टानादः। ॐ आगमार्थं तु देवानां गमनार्थं तु रक्षसां कुरु घण्टारवं तत्र देवताह्वानसूचकम्। ॐ उत्तप्तोज्ज्वलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकभित्तिका विलितैस्तम्भैः च हिमैः शुभैः मुक्ता जालविलम्ब्य वज्रैश्च सोपानकैः नानारत्नविनिर्मितैश्च कलशैरत्यन्तशोभावहं द्वारैश्चामररत्नराजगचितैः शोभावहैर्मण्डितं रत्नाग्र्यैरपि शङ्खपद्मधवलैः प्रभ्राजितं स्वस्तिकैः माणिक्योज्ज्वलदीपदीप्तिविलसल्लक्ष्मीविलासात्पदं ध्यायेन मण्डपमर्चनेषु सकलेष्वैवं विधं साधकः। मण्डपदेवताभ्यो नमः। सकलपूजार्थे गन्धाकृतपुष्पं समर्पयामि। भोदीप ब्रह्मरूपस्त्वं कर्मसाक्षी ह्यविघ्नकृतः यावत् कर्म समाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। दीपनाथाय नमः। सकलपूजार्थे गन्धाकृतपुष्पं समर्पयामि। कलशस्थापनार्थम् अभिमन्त्रणे विनियोगः। ॐ महीद्यो पृथिवी च नैमयन्यमिमिकृतां पिप्रतान्नो भरीमभिः ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै कृणोति ब्राह्मणत्वं राजन् पारयामसि। ॐ आकलशे धाविति पवित्रे परिषिच्यते उक्थैर्यज्ञेषु वर्धते। ॐ इमं मे गङ्गे मुने सरस्वती सुतो दृष्टुं तापरुण्या असिक्न्यमरुदुर्देवतस्तयार्जीकीये शृणुया व्योमया। ॐ गन्धद्वारां दुराधर्कां नित्यपुष्टाङ्गरेहिणीम् ईश्वरीं सर्वभूतानां तामिहोपभये श्रियम्। ॐ काण्डात् काण्डात् प्ररोहन्ति परुषः परुषः परे एवानो दूर्वे प्रतनु सहस्रेण शतेन च। ॐ अश्वत्थेवो निषदनं वर्णेवोऽवसरिकृता गोभाजेत् किलात्सयत्तन्वतपुरुषम्। ॐ या फलनीर्या अपरापुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वं हतः। ॐ सहि रत्नानि दाशुके स्वाति सविता भगाः तं भागं चित्रमीमहे। ॐ हिरण्यरूपस्य हिरण्यसमुद्रपार्वात्सेदु हिरण्यवर्णः हिरण्ययात् परियोनेर्षद्या हिरण्यदादत्यन्नमस्मै। ॐ युवासु वाता परिभीता आगात्सौ श्रेयान् भवति जायमानः तन्धीरासकवय उन्नयन्ति स्वाध्यो मनसा देवयन्ताः पूर्णादर्विपरापरथपूर्णापरापता वस्नेव विक्रीणावः ऊर्जं शतक्रतो। ॐ भूः वरुणं मावाहयामि भुवः वरुणं मावाहयामि स्वः वरुणं मावाहयामि भूर्भुवः स्वः वरुणं मावाहयामि। तत्त्वायामि शुनश्शेपो वरुणस्तृटुपकलशे वरुणावाहनि विनियोगः। ॐ तत्त्वायामि ब्रह्मणा वन्दमानः सदाशा तेजमानो हिर्भिः अहेळमानुर्णिह बुद्धिर्गं समानायुः प्रमुखीः। कलशे वरुणं साङ्गं सपरिवारं सायुधं सशक्तिकम् अत्रावाहयामि स्थापयामि पूजामि नमः। भो वरुण अत्रागच्छ हि दृष्टपूजां ग्रहण वरदो भव। जलाभिमन्त्रणे विनियोगः। ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे ददातना महेरणाय चक्षसे यो वशिवतमूर्तस्य भायतेनाः उषतिरिव मातराः तस्मा अरङ्गमामवाः यस्य क्षया जन्मथ आपो जनयथा जनः। ॐ न हि ते क्षत्रं न तहो न मन्युमयश्च नामि पतयन्त आपुः नेमा आपो निमिषञ्चरन्ति नैवा तस्य परिमिनन्त्यभ्वम्। अबुध्ने राजा अवरुणो वनस्योर्ध्वं स्तूपं ददते पूतदक्षः नीचीनास्तुरुपरि बुध्न येषामस्मे अन्तर्निहिता केतवस्युः। उर्विः राजा वरुणश्चकार सूर्याय पन्थामन्वेतवावो अपदे पादा प्रतिधातवे करुतापवक्ता हृदया विदश्च। प्रायश्चित ओम स्वादिष्टयामदिष्टया पवसोमधारया इंद्राय पातवे सुदः रक्षोहा विश्वचर्षिणिर्भयो नमयो हतं दुणासरस्थमासदत वरिवो धातमो भवमभीष्टो वृत्रहन्तमः पर्हिराधो मघोनाम् अभ्यर्घमहानां देवानामिति मन्धसा अभिवाजमुतश्रवाः त्वामच्छाचरामसि तदीर्थं दिवे दिवे इन्दो त्वेन आशताः पुनातीते परिसृतं सोमं सूर्यस्य दुहिता पारेण शश्वतात्ना तमिमणिमि समर्य आगृह्णन्ति योषाणो दश स्वसारः पार्ये दिवि तमिमिन्वन्त्यग्रुवो धमन्ति बाकुरनृतिं त्रिधातु वारणं मधो अभीमग्न्याउत शृणन्ति धेनवशिशुं सोममिन्द्राय पातवे अस्येदिन्द्रो मदेश्वा वृत्रा वृत्राणि जिघ्नते शूरो मघा च मुंहते अनेन जलाभिमन्त्रणेन जलान्तर्यामि वरुणप्रियतां कृष्णार्पणमस्तु। ब्रह्मादि सर्वतो भद्रमण्डलदेवतावाहन पूजनं करिष्ये। तण्डुलपुञ्जेषु ॐ भूर्भुवः स्वः ब्रह्मणे नमः। ॐ भूर्भुवः स्वः सोमाय नमः। ॐ भूर्भुवः स्वः ईशानाय नमः। ॐ भूर्भुवः स्वः इन्द्राय नमः। ॐ भूर्भुवः स्वः अग्नये नमः। ॐ भूर्भुवः स्वः यमाय नमः। ॐ भूर्भुवः स्वः निर्ऋतये नमः। ॐ भूर्भुवः स्वः वरुणाय नमः। ॐ भूर्भुवः स्वः वायवे नमः। ॐ भूर्भुवः स्वः अष्टवसुभ्यो नमः। ॐ भूर्भुवः स्वः एकादशरुद्रेभ्यो नमः। ॐ भूर्भुवः स्वः द्वादशादित्येभ्यो नमः। ॐ भूर्भुवः स्वः अश्विभ्यां नमः। ॐ भूर्भुवः स्वः विश्वेभ्यो देवेभ्यो नमः। ॐ भूर्भुवः स्वः सप्तयक्षेभ्यो नमः। ॐ भूर्भुवः स्वः सर्पेभ्यो नमः। ॐ भूर्भुवः स्वः गन्धर्वाप्सरोभ्यो नमः। ॐ भूर्भुवः स्वः स्कन्दाय नमः। ॐ भूर्भुवः स्वः नन्दीश्वराय नमः। ॐ भूर्भुवः स्वः शूलाय नमः। ॐ भूर्भुवः स्वः महाकालाय नमः। ॐ भूर्भुवः स्वः दक्षाय नमः। ॐ भूर्भुवः स्वः दुर्गायै नमः। ॐ भूर्भुवः स्वः विष्णवे नमः। ॐ भूर्भुवः स्वः स्वधायै नमः। ॐ भूर्भुवः स्वः मृत्युरोगेभ्यो नमः। ॐ भूर्भुवः स्वः गणपतये नमः। ॐ भूर्भुवः स्वः अद्भ्यो नमः। ॐ भूर्भुवः स्वः मरुद्भ्यो नमः। ॐ भूर्भुवः स्वः पृथिव्यै नमः। ॐ भूर्भुवः स्वः गङ्गादिसर्वनदीभ्यो नमः। ॐ भूर्भुवः स्वः सप्तसागरेभ्यो नमः। ॐ भूर्भुवः स्वः मेरवे नमः। ॐ भूर्भुवः स्वः गदायै नमः। ॐ भूर्भुवः स्वः त्रिशूलाय नमः। ॐ भूर्भुवः स्वः वज्राय नमः। ॐ भूर्भुवः स्वः शक्तये नमः। ॐ भूर्भुवः स्वः दण्डाय नमः। ॐ भूर्भुवः स्वः खड्गाय नमः। ॐ भूर्भुवः स्वः पाशाय नमः। ॐ भूर्भुवः स्वः अङ्कुशाय नमः। ॐ भूर्भुवः स्वः गौतमाय नमः। ॐ भूर्भुवः स्वः भरद्वाजाय नमः। ॐ भूर्भुवः स्वः विश्वामित्राय नमः। ॐ भूर्भुवः स्वः कश्यपाय नमः। ॐ भूर्भुवः स्वः जमदग्नये नमः। ॐ भूर्भुवः स्वः वसिष्ठाय नमः। ॐ भूर्भुवः स्वः अरुन्धत्यै नमः। पूर्वादिक्रमेण ॐ भूर्भुवः स्वः ऐन्द्रियै नमः। ॐ भूर्भुवः स्वः कौमार्यै नमः। ॐ भूर्भुवः स्वः ब्राह्म्यै नमः। ॐ भूर्भुवः स्वः वाराह्यै नमः। ॐ भूर्भुवः स्वः चामुण्डायै नमः। ॐ भूर्भुवः स्वः वैष्णव्यै नमः। ॐ भूर्भुवः स्वः माहेश्वर्यै नमः। ॐ भूर्भुवः स्वः वैनायक्यै नमः। ॐ ग्रहा वै प्रतिष्ठा सूक्तं तत्प्रतिष्ठितमया वाचा शंस्तव्यं तस्माद्यद्यपि दूर्वपशून् लभते ग्रहानेवे नानाजिगमिषति ग्रहा हि पशूनां प्रतिष्ठा प्रतिष्ठा सुप्रतिष्ठितमस्तु। ब्रह्मज्ञानं प्रथमं पुरस्ताभिसीमतसृचो वेन आवह सबुध्न्या उपमा अस्य विष्टा सतश्च योनिमसतश्च विवाह। ब्रह्मादि सर्वतो भद्रमण्डलदेवताभ्यो नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि। देवस्य मुखमारभ्य दिशं प्राचीं प्रकल्पयेत तदादिपरिवाराणां अङ्गाद्यावरणस्थिति पीठपूजां करिष्ये। हस्ते पुष्पाक्षतान् पुष्प्यं तुलसीदलं हस्ते गृहीत्वा करौ सम्पुटीकृत्य ॐ ॐ नमो नारायणाय ॐ ॐ पम्परदेवतायै नमः। गुङ्गुरुभ्यो नमः। दक्षिणें सं सर्वदेवताभ्यो नमः। पुनः सव्यं सं सर्वगुरुभ्यो नमः। आग्नेयादिकोणेषु पादादो भागे ॐ गङ्गरुडाय नमः। ॐ वें वेदव्यासाय नमः। दुन्दुर्गायै नमः। ॐ सं सरस्वत्यै नमः। ॐ धर्म सं सरस्वत्यै नमः। पादोर्ध्वभागे तेषु कोणेषु धर्माधिपते ॐ ययमाय नमः। ज्ञानाधिपतये वां वायवे नमः। वैराग्याधिपतये ॐ शिं शिवाय नमः। ॐ ऐश्वर्याधिपतये इं इन्द्राय नमः। अधर्माधिपतये निन्निरतये नमः। ज्ञानाधिपतये दुन्दुर्गायै नमः। ॐ अवैराग्याधिपतये काङ्कामाय नमः। ॐ मनेश्वर्याधिपतये ॐ रुं रुद्राय नमः। पीठादो मध्यभागे ॐ पं परमपुरुषाय नमः। आधाररूपिण्यै ॐ शं शक्त्यै नमः। ॐ वां वायुकूर्माय नमः। ॐ अं अनन्ताय नमः। ॐ ब्रह्मपृथिव्यै नमः। ॐ क्षीं क्षीरसागराय नमः। ॐ श्वें श्वेतद्वीपाय नमः। ॐ दिव्यरत्नात्मकमहामण्डपाय नमः। ॐ ओं पं पद्माय नमः षट्कोणपद्मं ध्यात्वा सूर्यमण्डले नान्नारायणाय नमः तदुपरि सोममण्डले विष्णवे नमः उताशनमण्डले नान्नारसिंहाय नमः देवस्य सव्ये संसत्त्वाभिमानिन्यै श्रीं श्रियै नमः रजोभिमानिन्यै भूं भूम्यै नमः तमोभिमानिन्यै दुन्दुर्गायै नमः पूर्वार्कसोपानेषु ओं आमात्मने नमः ओं मं मन्त्रात्मने नमः ओं पं परमात्मने नमः ओं ज्ञां ज्ञानात्मने नमः ओं विं विमलायै नमः ओं मुं उत्कर्षण्यै नमः ओं ज्ञां ज्ञानायै नमः ओं क्रीं क्रियायै नमः ओं यों योगायै नमः ओं प्रं प्रंशै नमः ओं संसत्यायै नमः ओं ईं ईशानायै नमः ओं अं अनुग्रहायै नमः तदुपरि योगपीठस्वरूपात्मने अं अनन्ताय नमः विष्णोराचनभूताय दिव्यरत्नमयाय च प्रधानपुरुषेशाय महापीठाय ते नमः। पीठदेवताः आवाह्य आसनादिकं देवेन सह दद्यात्। स्थापितकलशे ओं भूः महाविष्णुं आवाहयामि भुवः महाविष्णुं स्वः महाविष्णुं भूर्भुवः स्वः महाविष्णुं आवाहयामि। अस्य श्रीनारायणाष्टाग्रमन्त्रस्य अन्तर्यामि दैवी गायत्रिन्दः श्रीमाल महाविष्णुवावाहने नियोगः इदं विष्णुः काणो मे धातिर्विष्णुर्गायत्री विष्णुवावाहने नियोगः। ओम ओम नमो नारायणाय ओम ओम इदं विष्णुरुचक्रमे त्रेधानि दधे पदं समूढमस्य पांसुरे। ओम ओम नमो नारायणाय ओम मुख्यप्राणान्तर्गत श्रीमहाविष्णुं साङ्गं सपरिवारं सायुधं सशक्तिकम् अत्र आवाहयामि स्थापयामि पूजयामि नमः। भो महाविष्णो अत्रागच्छ यः तिष्ठ पूजां ग्रहणवरदो भव। ओम भूर्भुवः स्वः विनायकाय नमः। ओं भूर्भुवः स्वः दुर्गायै नमः। ओं भूर्भुवः स्वः क्षेत्रपालाय नमः। ओं भूर्भुवः स्वः वायवे नमः। ओं भूर्भुवः स्वः अन्तरिक्षाय नमः। ओं भूर्भुवः स्वः अश्विभ्यां नमः। पूर्वादि ओं भूर्भुवः स्वः इन्द्राय नमः। ओं भूर्भुवः स्वः अग्नये नमः। ओं भूर्भुवः स्वः यमाय नमः। ओं भूर्भुवः स्वः निर्ऋतये नमः। ओं भूर्भुवः स्वः वरुणाय नमः। ओं भूर्भुवः स्वः वायवे नमः। ओं भूर्भुवः स्वः सोमाय नमः। ओं भूर्भुवः स्वः ईशानाय नमः। ओं तदस्तु मित्रावरुणा तदग्ने संयोरस्मभ्यमिदमस्तु शस्तम् अशीमहि गादमत प्रतिष्ठां नमो दिवे बृहते साधनाय ग्रहा वै प्रतिष्ठा सूक्तं तत्प्रतिष्ठितमया वाचा संस्तव्यं तस्माद्यद्यपि दूर्वपशून् लभते ग्रहानेवे नानाजिगमिषति ग्रहा हि पशूनां प्रतिष्ठा प्रतिष्ठा सुप्रतिष्ठितमस्तु। आवाहित श्री महाविष्णुप्रीत्यर्थं ध्यान आवाहनादि षोडशोपचार पूजनं च करिष्ये। अथ ध्यानम् उद्यद्भास्वसमाभासश्चिदानन्दैकदेहवान् चक्रशङ्खगदापद्मधरोऽध्येयोऽहमीश्वरः लक्ष्मीधराभ्यां माश्लिष्टस्वमूर्तिगणमध्यगः ब्रह्मवायुशिवायीश विपैश्चक्रादिकैरपि सेव्यमानोऽधिकं भक्त्या नित्यनिःशेषशक्तिमान् मूर्तयुष्टापि ध्येयाश्चक्रशङ्खवराभयैः युक्ताः प्रदीपवर्णाश्च सर्वाभरणभूषिताः। ओं ओं नमो नारायणाय श्रीमहाविष्णवे नमः। ध्यायामि ध्यानं समर्पयामि। ओं सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपात स भूमिं विश्वतो वृत्वात्यतिष्ठद्दशाङ्गुलम्। ओं ओं नमो नारायणाय ओं महाविष्णवे नमः। आवाहनं समर्पयामि। आवाहितो भव संस्थापितो भव सन्निहितो भव सन्निरुद्धो भव सन्मुखो भव अवगुण्ठितो भव पूजाङ्ग्रहाण प्रसीद प्रसीद। आवाहनं समर्पयामि। ओं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानो यदन्येनातिरोहति। ओं ओं नमो नारायणाय महाविष्णवे नमः। आसनं समर्पयामि। सान्निध्यार्थे न्यासांश्च करिष्ये। ओं ओं नमो नारायणाय ओं ओं नमो नारायणाय ओं ओं नमो नारायणाय ओं ओं भूः अग्न्यात्मने अनिरुद्धाय हृदयाय नमः। ओं भुवः वायुवात्मने प्रद्युम्नाय हृदये स्वाहा। ओं स्वाहा सूर्यात्मने संकर्षणाय शिखाभूषण। ओं भूर्भुवः स्वाहा प्रजापत्यात्मने वासुदेवाय कवचाय हुम्। ओं सत्यं नारायणाय अस्त्राय फट। एतेषां मातृकामन्त्राणाम् अन्तर्यामि ऋषि शिरसि दैवी गायत्री छन्दः मुखे अजातिरूपेषु लक्ष्मीनारायणो देवता हृदये जपे विनियोगः। अथ ध्यानम् उद्यद्भास्वसमाभासच्चिदानन्देकदेहवान् चक्रशङ्खगदापद्मधरोऽध्येयोऽहमीश्वरः लक्ष्मीधराभ्यामाश्लिष्टसुमूर्तिगणमध्यगः ब्रह्मवायुशिवाहीश विपैश्चक्रादिकैरपि सेव्यमानोऽधिकं भक्त्या नित्यनिःशेषशक्तिमान् मूर्तयोष्टापिध्येयाश्चक्रशङ्खवराभयैः। ओं तादृग्रूपा च पञ्चाशत् ज्ञानमुद्राभयोदिताः टङ्की दण्डी च धन्वी च तत्तद्युक्ता त्वामतः ध्यायेन्द्रसिंहमरुत्रवेतनेतं जानुप्रसक्तकरैर्ममधाभराभ्यां चक्रन्दरं च दधतं प्रियया समेतं दिग्मां कोट्यधिक तेज समग्र शक्तिं अजादिरूपी लक्ष्मीनारायण प्रेरणया अजादिरूपी लक्ष्मीनारायण प्रीत्यर्थं मात्रकान्यासं करिष्ये। ओम अम्मजाय नमः शिरसे, ओम आमानन्दाय नमः सर्वस्मिन् मुखे, इं इन्द्राय नमः दक्षिणनेत्रे, ईं ईशाय नमः वामनेत्रे, ऊं उग्राय नमः दक्षिणकर्णे, ओम ऊं ऊर्जाय नमः वामकर्णे, ऋं ऋतुम्राय नमः दक्षिणनासापुटे, ऋं ऋघामे वामनासापुटे, ओम द्रं दृक्षाय नमः दक्षिणकपोले, नृं नृजय नमः वामकपोले, ऐं एकात्मे नमः ऊर्ध्वोष्ठे, ओम ऐं ऐं राम रुद्रोष्ठे, ओम ओजोपते नमः ऊर्ध्वदन्तपङ्क्तौ, ओम औं औरसाय नमः अधोदन्तपङ्क्तौ, ओम अं अन्ताय नमः मूर्ध्ने, ओम अः अर्धगर्भाय नमः वाचि, दक्षिणबाहुसन्धिचरक्षय अग्रे च, ओम गङ्गपिलाय नमः गङ्गपतये नमः गङ्गरुडासनाय नमः गङ्घर्माय नमः गङ्गसाराय नमः वामबाहुसन्धिचतुष्टय अग्रे च, ओम चञ्चारमङ्गाय नमः छन्दोगम्याय नमः, ओम जञ्जनार्दनाय नमः, ओम झञ्झाटितारे नमः, ओम ञञ्जमाय नमः दक्षिणपारिसन्धिष्वग्रे च, ओम टण्टङ्किने नमः ठण्ठलकाय नमः डण्डरकाय नमः ढण्ढरिणे नमः, ओम नन्नात्मने नमः वामपादसन्धिष्वग्रे च, ओम दन्ताराय नमः ओम थन्थपाय नमः, ओम दन्दण्डिने नमः धन्धन्विने नमः नन्दम्याय नमः, ओम पंपराय नमः दक्षिणकुक्षो भम्बलिने नमः वामकुक्षो भम्बलिने नमः पृष्ठे, ओम भम्भगाय नमः गुह्ये, ओम मम्मनवे नमः तुन्दे, ओम यं यज्ञाय नमः हृदये, ओम रं रामाय नमः त्वचीलं लक्ष्मीपतये नमः चर्मणि, ओम मम्मराय नमः मांसे, शं शान्तसंविदे नमः रुधिरे, ओम शं षड्गुणाय नमः मेरसे, ओम संसारात्मने नमः मज्जायां हं हंसाय नमः अस्थिसन्धिषु, ओम लम्लालुकाय नमः प्राणे, क्षं नृसिंहाय नमः लक्ष्मी नृसिंहाय नमः जीवे मात्रकान्यासेन भगवान् श्रीलक्ष्मीनारायण प्रियतां प्रीतो भवतु। तत्सत् श्रीकृष्णार्पणमस्तु। ओम ओम नमो नारायणाय, ओम नमो नारायणाय, ओम नमो नारायणाय, ओम ओम भूः अग्न्यात्मने अनिरुद्धाय हृदयाय नमः, भुवः वायुवात्मने वृद्धिम्नाय हृदये स्वाहा, ओम स्वाहा सूर्यात्मने संकर्षणाय शिखावृढ, ओम भूर्भुवः स्वः प्रजापत्यात्मने वासुदेवाय कवचाय हुम सत्यं नारायणाय अस्त्राय फट। एतेषां तत्त्वमन्त्राणाम् अन्तर्यामि ऋषि शिरसे दैवी गायत्री छन्दः मुखे शक्त्यादि तत्त्वरूपे श्रीलक्ष्मीनारायणो देवता तत्त्वन्यासे विनियोगः प्रधानोपमवर्णानि द्विभुजान्यप्यशेषतः कृताञ्जलिपुटान्येव प्रधानन्तं हरिं प्रति तत्त्वान्तर्यामि लक्ष्मीनारायण प्रेरणया तत्त्वान्तर्लक्ष्मीनारायण प्रीत्यर्थं तत्त्वन्यासे विनियोगः। ओम प्राय शक्त्यात्मने च लक्ष्मीनारायणाभ्यां नमः, ओम प्राय प्रतिष्ठात्मने च लक्ष्मीनारायणाभ्यां नमः, ओम प्राय संविदात्मने च लक्ष्मीनारायणाभ्यां नमः, ओम प्राय स्फूर्त्यात्मने च लक्ष्मीनारायणाभ्यां नमः, ओम प्राय प्रवृत्त्यात्मने च लक्ष्मीनारायणाभ्यां नमः, ओम प्राय कलात्मने च लक्ष्मीनारायणाभ्यां नमः, ओम प्राय विद्यात्मने च लक्ष्मीनारायणाभ्यां नमः, ओम प्राय मत्यात्मने च लक्ष्मीनारायणाभ्यां नमः, ओम प्राय नियत्यात्मने च लक्ष्मीनारायणाभ्यां नमः, ओम प्राय मायात्मने च लक्ष्मीनारायणाभ्यां नमः, ओम प्राय कालात्मने च लक्ष्मीनारायणाभ्यां नमः, ओम पराय पुरुषात्मने ब्रह्मवायुभ्यां नमः इति मालाकारेण न्यसेत हृदये। ओम पराय अव्यक्तात्मने ब्रह्माणि भारतीभ्यां दक्षिणबाहो, ओम पराय महदात्मने ब्रह्मवायुभ्यां वामबाहो, ओम पराय अहंकारात्मने गरुडशेषरुद्रेभ्यं दक्षिणोरौ, ओम पराय मनात्मने स्कन्देन्द्राभ्यां नमः वामोरौ ततो दक्षिणहस्ताङ्गुष्ठादि पञ्चाङ्गुलेषु, ओम पराय श्रोत्रात्मने दिग्देवताभ्यां, ओम पराय त्वगात्मने प्राणाय नमः, ओम पराय चक्षुरात्मने सूर्याय नमः, ओम पराय जिह्वात्मने वरुणाय नमः, ओम पराय घ्राणात्मने अश्विभ्यां नमः वामहस्ताङ्गुष्ठादि पञ्चाङ्गुलेषु, ओम प्राय वागात्मने वह्नये नमः, पाय पाण्यात्मने दक्षाय नमः, ओम प्राय पादात्मने जयन्ताय नमः, ओम प्राय पायवात्मने मित्राय नमः, ओम प्राय उपस्थात्मने मनवे नमः ततो दक्षिणपादाङ्गुष्ठादि पञ्चाङ्गुलेषु, ओम प्राय शब्दात्मने बृहत्परिप्राणाभ्यां नमः, ओम प्राय स्पर्शात्मने अपानाय नमः, ओम प्राय रूपात्मने व्यानाय नमः, ओम प्राय रसात्मने उदानाय नमः, ओम प्राय गन्धात्मने समानाय नमः ततो वामपादाङ्गुष्ठादि पञ्चाङ्गुलेषु, ओम प्राय आकाशात्मने महागणपतये नमः, ओम प्राय वायुवात्मने वायवे नमः, ओम प्राय तेजात्मने वह्नये नमः, ओम प्राय अवात्मने वरुणाय नमः, ओम प्राय पृथिव्यात्मने शनैश्चरद्राभ्यां नमः। अनेन तत्त्वन्यासेन भगवान् तेन श्रीलक्ष्मीनारायण प्रियतां तत्सत् श्रीकृष्णार्पणमस्तु। ओम ओम नमो नारायणाय ओम इति मूलेन प्राणायामः। ओम ओम विश्वाय नमः शिरसि नन्तैसान्यनेत्रयोः, ओम प्राज्ञान मनासायान्वान् तुर्यान् महावाची रामात्मने हृदि यम अंतरात्मने नाभौ नाम परमात्मने जान्मोह यम ज्ञानात्मने पादयोः। ओम ओम क्रुद्धोल्काय हृदयाय नमः, महोल्काय हृदये स्वाहा, वीरोल्काय शिखाय उष्णदुल्काय कवचाय हुम सहस्रोल्काय स्त्राय फट। अस्य श्रीनारायणाष्टाक्रमन्त्रस्य अन्तर्यामि ऋषि शिरसि देवी गायत्री छन्दामुखे सवितृ श्रीलक्ष्मीनारायणो देवता हृदये जपे विनियोगः। ओम उद्यद्भास्वत्समाभासच्चिदानन्देकदेहवान् चक्र शङ्ख गदा पद्मधरोध्ये योहमेश्वरः लक्ष्मीधराभ्यामादिष्टसुमूर्तिगणमध्यगः ब्रह्मवायु शिवायिष विपैशक्रादिकैरपि सेव्यमानोऽधिकं भक्त्या नित्यनिशेषशक्तिमान् मूर्तयोष्टाभिध्येयाश्चक्रशङ्कवराभयैः युक्ताः प्रदीपवर्णाश्च सर्वाभरणभूषिताः कलशे सान्निध्यार्थे 28वारं मूलमन्त्रजपं करिष्ये। ओम सानिध्यं कुरु देवेश सर्वसम्पत्करो मम विभो सकललोक। ओम नानी करता। ओम सानिध्यं कुरु देवेश सर्वसम्पत्करो मम विभो सकललोकेश कृष्ण विष्णो हरे प्रभो त्वां भक्त्या पूजयाम्यद्य भोगैर्घ्यादिविक्रमात्। अमुकमात्र ओम यागावसामकमात्र एवं यागावसानपर्यन्तम् अत्र स्थित्वा जनार्दन भक्तस्य मम पूजां त्वं गृहीत्वा पाहि मां प्रभो। नारायण नमस्ते तु प्रणतार्तिप्रणाशनं प्रसन्नो भव मे नित्यं कृपया भक्तवत्सल। आयुधान्याभरणादीन् विसृज्य स्नानार्थं मज्जनसनमागच्छेति विज्ञाप्य ॐ भद्रं कर्णैः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वां सत्तनूभिर्व्यशेम देवहितं यदायुः। ॐ इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्य पांसु। ॐ एतावानस्य महिमा तोज्यायांश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि। ॐ आपोहिष्टामयो भुवस्तान ऊर्ध्वे ददातना महेरणाय चक्षसे। ॐ ॐ नमो नारायणाय। ॐ महाविष्णवे महालक्ष्मी हस्तेन अर्घ्यं समर्पयामि। ॐ त्रिपादूर्ध्वौदयत्पुरुषः पादोऽस्यः भवत्मनाः ततो विश्वं व्यक्रामत्साशनानचनेभिः। ॐ अस्मिन् राष्ट्रे श्रियमावेशयाम्यतो देवी प्रतिपश्याम्यापः दक्षिणं पादमवने निजैस्मिन् राष्ट्रे इन्द्रियं दधामि। ॐ ॐ नमो नारायणाय महाविष्णवे महासरस्वती हस्तेन पाद्यं समर्पयामि। ॐ तस्माद् विराड जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः। ॐ शन्नो देवीरभिष्ट आपो भवन्तु पीतये संयोरभिद्रवन्तु नः। ॐ ॐ नमो नारायणाय महाविष्णवे महारति हस्तेन आचमनं समर्पयामि। माध्वीर्न सन्तोषधीः मधुनक्तमधो माध्वीर्न सन्तोषधीः। ॐ ॐ नमो नारायणाय पितामहहस्तेन मधुपर्कं समर्पयामि। ॐ नमो नारायणाय शान्तिहस्तेन पुनराचमनं समर्पयामि। ॐ यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मचरद्धभिः। ॐ आप्याय स्वतमेरुते विश्वदा सोमवृष्ण्यं भवावाजस्य सङ्गधे पयस्नानं समर्पयामि। पयस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि। ॐ दधिक्रावणोकार जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत् प्रणायुहितार्हत दधिस्नानं समर्पयामि। शुद्धोदकस्नानं समर्पयामि। ॐ घृतं मिमिक्ष्वे घृतमस्य योनिर्घृते श्रितो घृतमस्य धाम अनुष्वधमावहमादय स्वस्वाहा घृतं ऋषिमख्य हव्यं घृतस्नानं समर्पयामि। घृतस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि। ॐ मधुवातारताय ते मधुक्षरन्ति सिन्धवः माध्वीर्न सन्त्वोषधीः मधुनक्तमुतोषति मधुमत्पार्थिवं रजाः मधुद्यौर स्तुनः पिता मधुमान्नो वनस्पतिर्मधुमावस्तु सूर्याः माध्वीर्गावो भवन्तु नः। ॐ ॐ नमो नारायणाय मधुस्नानं समर्पयामि। शुद्धोदकस्नानं समर्पयामि। ॐ स्वादुराय हवितु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमावदाभ्यः। ॐ ॐ नमो नारायणाय। ॐ आवाहितदेवताः सह महाविष्णवे नमः। गुडस्नानं समर्पयामि। गुडस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि। कलशोदकेन ॐ आपो हिष्टामयो भुवस्तान ऊर्ध्वे महेन्द्राय चक्षसे योगशिवतमोरसस्य भाये देहनः सुखतीर्योमाः तस्मात् ओम नारायणाय ओम महाविष्णवे महाविष्णु समर्पयामि स्नानानन्तरे आचमनं समर्पयामि। ओम सुप्रतिष्ठितमस्तु। ॐ तन्यज्ञं बर्हिः प्रोक्षं पुरुषं जातमवन्तः तेन देवा अयजन्त साध्यार्भयश्चये। ॐ इमं वस्त्राणि पीवसारो साधैवो रचिद्रामुतौ हसनाः अवादितमलोकान् विश्वरतेन मित्रावरुणासतेथे। ॐ नारायणाय ॐ वस्त्रयुग्मं समर्पयामि आत्मनाथे जन्म दत्त्वा। ॐ नारायणाय ॐ किरीटादिभूषणं समर्पयामि तुलसीं दत्त्वा। ॐ तस्मात् यज्ञात् बहुप्रसंहृतं हृदाद्यं पशून्तामुष्टप्रेवाय व्यानारण्यान् धान्याश्चये। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापते यत् सहजं पुरस्तात् आदित्यमग्र्यं शुभ्रं यज्ञोपवीतं परमस्तु तेनः। ॐ नारायणाय ॐ यज्ञोपवीतं यज्ञोपवीतयुग्मं समर्पयामि आत्मनाथे जन्म दत्त्वा। ॐ तुलसीकृतानुदानो पूजयित्वा पञ्चभिर्रचिता माला वैजयन्ती गच्छते। ॐ नारायणाय वैजयन्ती मालार्थे तुलसीदलं समर्पयामि भोगसिंहासनमागच्छेत्यात्मं दत्त्वा। ॐ तस्मात् यज्ञात् बहुसर्गस्सामायजग्रे छन्दांसि जग्रे तस्मात् यजुस्तस्मात् जायत श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं मनोहरं विलेपनं श्रेष्ठं प्रीत्यर्थं विधिहनाम्। ॐ गन्धर्वारान्तराधर्गां नित्यपुष्टां करीषिमयीम् ईश्वरीं सर्वभूतानां काम्यभोगभयेन्द्रियम्। ॐ नारायणाय ॐ श्रीमहाविष्णवे महागन्धं समर्पयामि। ॐ तस्मात् शिवाय जायन्ते तेजो भयादरः राहोभयन्ते तस्मात् तस्मात् जाताः जातयाः माल्यादिगम्भीरे मालत्यादीनि वै प्रभो भयार्तानि पूजार्थं पुष्पाणि विदधीहताम्। ॐ याः परिणीयाः पराः पुष्पायाश्च पुष्पिणीः बृहस्पतिभूतास्तावं जन्मोहरतः। ॐ नारायणाय ॐ महाविष्णवे महापुष्पं समर्पयामि देवस्य सन्ध्यां कालयित्वा फूल तुलसी ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। इदमर्घ्यं दत्तं मम। ओम चण्डाभिमानिन्ये दुर्गायै नमः, चण्डाभिमानिन्ये श्रीशिवाय नमः, जलाभिमानिन्ये कामायै नमः, पद्माभिमानिन्ये ओम भूभूम्यै नमः, धर्माभिमानिन्ये ओम दुर्गायै नमः, खड्गाभिमानिन्ये ओम विद्यायै नमः, शारदाभिमानिन्ये ओम संसरस्वत्यै नमः, बाणाभिमानिन्ये ओम दुर्गात्मकप्राणाय नमः, ओम श्री सत्ताभिमानिन्ये लक्ष्म्यै नमः, वनमालात्मिकायै ओम श्रीं शिवाय नमः, कुशलाभिमानिन्ये ओम श्रीं शेषाय नमः। इति सम्पूज्य देवस्य आवरणपूजां करिष्ये। मध्ये ओम श्री नारायणाय नमः। देवस्य वामपार्श्वस्थितायै सुवर्णवर्णायै सुकुलवसनायै विचित्राभरणभूषितायै ब्रह्महस्तायै धर्मकन्यसरोजिनायै ओम लक्ष्म्यै नमः। ओम देवस्य दक्षिणपार्श्वस्थितायै दुर्वादशान्तायै विचित्राभरणभूषितायै धर्मकन्यसरोजिनायै ओम धनधरायै नमः। प्रथमावरणपूजां समर्पयामि। पूर्वादितो। देवेभ्यो ओम कृतघोरकाय नमः ओम महोरकाय नमः ओम वीरोरकाय नमः ओम विद्युताय नमः आग्नेयादिगुणेभ्यो ओम संग्रहघोरकाय नमः ओम संग्रहघोरकाय नमः ओम संग्रहघोरकाय नमः ओम संग्रहघोरकाय नमः इति द्वितीयावरणं समर्पयामि। पूर्वादिगुणेभ्यो ओम वासुदेवाय नमः ओम संग्रहाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः आग्नेयादिगुणेभ्यो ओम मायायै नमः ओम चन्द्रायै नमः ओम कृष्णायै नमः ओम शां शान्त्यै नमः तृतीयावरणं समर्पयामि। पूर्वादिचतुर्भ्यो गुणेषु एकम् ओम क्लीं केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम विष्णवे नमः ओम मरुदेवाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्री श्रीधराय नमः ओम ब्रह्मविद्येशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः चतुर्थावरण पूजां समर्पयामि। पूर्वादिचतुर्भ्यो गुणेषु एकम् ओम मत्स्याय नमः ओम पूर्णाय नमः ओम हराय नमः ओम नारायणाय नमः ओम वामनाय नमः ओम भागवाय नमः ओम रामाय नमः ओम कृष्णाय नमः ओम बुद्धाय नमः ओम गंगर्भे नमः ओम अनंताय नमः ओम विश्वरूपाय नमः पंचमावरण पूजां समर्पयामि। पूर्वादिचतुर्भ्यो ओम अनंताय नमः ओम ब्रह्मणे नमः ओम वाम वायुवे नमः ओम ईशानाय नमः आग्नेयादिगुणेषु वाम वारुणे नमः ओम गायत्र्यै नमः ओम भां भारत्यै नमः ओम गिरिजाय नमः देवस्याग्रे ओम गंगरुणाय नमः तत्वामपार्श्वे ओम सौं सौधर्म्यै नमः षष्ठावरण पूजां समर्पयामि। पूर्वादिचतुर्भ्यो ओम इंद्राय नमः ओम अग्नये नमः ओम यज्ञाय नमः ओम निरतये नमः ओम गंगरुणाय नमः ओम वाम वायुवे नमः ओम सोम सोमाय नमः ओम ईशानाय नमः निरद्वैर्णय मध्ये ओम अनंताय नमः ईशेन्द्रियोर मध्ये ब्रह्मणे नमः इति सप्तमावरण पूजां समर्पयामि। आवरणदेवताभ्यो नमः दशोपचारार्थे गन्धात्मकपुष्पं समर्पयामि। आवरणपूजनेन भगवान् महाविष्णु प्रीयतां तत्सर्वं कृष्णार्पणमस्तु। यजमान अंगुठानो कलशाला घेते पूजे यजमान आणि यजमान आपो ज्योतिरसोमृतं ब्रह्म भूर्भुवस्वरोम देवतानां प्रीत्यर्थं प्रसन्न पूजनं च करिष्ये। तुम्ही संकल्प केलं तसं लघु विष्णूंच प्रधान कलशतो महाविष्णू। ओम अथ ध्यानम उद्यदादित्य संकाशं पीतवाससमच्युतं शङ्खचक्रगदापाणिं ध्यायेल्लक्ष्मीपतिं हरिं। ओम ओं नमो नारायणाय ओम महाविष्णवे नमः। ध्यायामि ओम श्रीखंडं चंदनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ प्रिय प्रीत्यर्थं प्रतिगृह्य समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पूजार्थं पुष्पाणि पुष्पं समर्पयामि। अष्टोत्तरशतनाम पूजनं च करिष्ये। दारल्यांनी ओम म्हणचे, बायलांनी श्री म्हणचे। ओम श्रीकृष्णाय नमः। ओम केशवाय नमः। ओम केशिशत्रवे नमः। ओम सनातनाय नमः। ओम कंसारये नमः। ओम धेनुकारये नमः। ओम शिशुपालरिपवे नमः। ओम यशोदानंदनाय नमः। ओम प्रभवे नमः। ओम शौरये नमः। ओम पुंडरीकनिभेक्षणाय नमः। ओम दामोदराय नमः। ओम जगन्नाथाय नमः। ओम जगत्कर्त्रे नमः। ओम जगत्प्रियाय नमः। ओम नारायणाय नमः। ओम बलिध्वंसिने नमः। ओम वामनाय नमः। ओम अदितिनंदनाय नमः। ओम विष्णवे नमः। ओम यदुकुलश्रेष्ठाय नमः। ओम वासुदेवाय नमः। ओम वसुप्रदाय नमः। ओम अनंताय नमः। ओम कैटभारये नमः। ओम मल्लजिते नमः। ओम नरकांतकाय नमः। ओम अच्युताय नमः। ओम श्रीधराय नमः। ओम श्रीमते नमः। ओम श्रीपतये नमः। ओम पुरुषोत्तमाय नमः। ओम गोविंदाय नमः। ओम वनमालिने नमः। ओम ऋषिकेशाय नमः। ओम अखिलार्तिघ्ने नमः। ओम नृसिंहाय नमः। ओम दैत्यशत्रवे नमः। ओम मत्स्यदेवाय नमः। ओम जगन्मयाय नमः। ओम भूमिधारिणे नमः। ओम महाकूर्माय नमः। ओम वराहाय नमः। ओम पृथ्वीपतये नमः। ओम वैकुंठाय नमः। ॐ पीतवाससे नमः। ॐ चक्रपाणये नमः। ॐ गदाधराय नमः। ॐ शङ्खभृते नमः। ॐ पद्मपाणये नमः। ॐ नन्दकिने नमः। ॐ गरुडध्वजाय नमः। ॐ चतुर्भुजाय नमः। ॐ महासत्त्वाय नमः। ॐ महाबुद्धये नमः। ॐ महाभुजाय नमः। ॐ महोत्सवाय नमः। ॐ महातेजसे नमः। ॐ महाबाहुप्रियाय नमः। ॐ प्रभवे नमः। ॐ विश्वक्सेनाय नमः। ॐ शार्गिणे नमः। ॐ पद्मनाभाय नमः। ॐ जनार्दनाय नमः। ॐ तुलसीवल्लभाय नमः। ॐ अपराय नमः। ॐ परेशाय नमः। ॐ परमेश्वराय नमः। ॐ परमक्लेशहारिणे नमः। ॐ परत्र सुखदाय नमः। ॐ परस्मयी नमः। ॐ हृदयस्थाय नमः। ॐ अम्बरस्थाय नमः। ॐ आर्याय नमः। ॐ मोहदाय नमः। ॐ मोहनाशनाय नमः। ॐ समस्तपातकध्वंसिने नमः। ॐ महाबलबलान्तकाय नमः। ॐ रुक्मिणीरमणाय नमः। ॐ रुक्मिणी प्रतिज्ञाखण्डनाय नमः। ॐ महते नमः। ॐ दामबद्धाय नमः। ॐ क्लेशहारिणे नमः। ॐ गोवर्धनधराय नमः। ॐ हरये नमः। ॐ पूतनारये नमः। ॐ मुष्टिकारये नमः। ॐ यमलार्जुनभञ्जनाय नमः। ॐ उपेन्द्राय नमः। ॐ विश्वमूर्तये नमः। ॐ व्योमपादाय नमः। ॐ सनातनाय नमः। ॐ परमात्मने नमः। ॐ परब्रह्मणे नमः। ॐ प्रणतार्तिविनाशनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ महामायाय नमः। ॐ योगविदे नमः। ॐ विष्टरश्रवसे नमः। ॐ श्रीनिधये नमः। ॐ श्रीनिवासाय नमः। ॐ यज्ञभोक्त्रे नमः। ॐ सुखप्रदाय नमः। ॐ यज्ञेश्वराय नमः। ॐ रावणारये नमः। ॐ प्रलम्भघ्नाय नमः। ॐ अक्षयाय नमः। ॐ अव्ययाय नमः। ॐ श्रीकेशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। गोविन्दाय नमः। ॐ विष्णवे नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ दामोदराय नमः। ॐ सङ्कर्षणाय नमः। ॐ वासुदेवाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अनिरुद्धाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ अधोक्षजाय नमः। ॐ नारसिंहाय नमः। ॐ अच्युताय नमः। ॐ जनार्दनाय नमः। ॐ उपेन्द्राय नमः। ॐ हरये नमः। ॐ श्रीकृष्णाय नमः। ॐ मत्स्याय नमः। ॐ कूर्माय नमः। ॐ वराहाय नमः। ॐ नारसिंहाय नमः। ॐ वामनाय नमः। ॐ भार्गवाय नमः। ॐ राघवाय नमः। ॐ कृष्णाय नमः। ॐ बुद्धाय नमः। ॐ कल्किने नमः। ॐ अनन्ताय नमः। ॐ विश्वरूपाय नमः। अनेन विष्णु अष्टोत्तरशतनामभिः केशवादि चतुर्विंशतिनामभिः मत्स्यादि दशनामभिश्च तुलसीदलसमर्पणेन भगवान् महाविष्णुप्रियतां प्रीतो भवतु। तत्सत् श्रीकृष्णार्पणमस्तु। धूपाद्युपचारपूजनं च करिष्ये। ॐ यत्पुरुषं यदधुः कल्पयन् मुखं किमस्य को बाहू का ऊरुपादा उच्येते। ॐ वनस्पत्युद्भो धूपो गन्धाढ्यो गन्धोत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। ॐ ॐ नमो नारायणाय महाविष्णवे नमः धूपमाघ्रापयामि। ॐ तयसां ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत साज्यं त्रिवर्तसंयुक्तं वह्निना योजितं मया दीपं ग्रहाण देवेश त्रैलोक्यतिमिरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाद्घोरा दीपज्योतिर्नमोऽस्तु ते। धूपदीपौ समर्पयामि। नैवेद्यार्थे स्थापित देवस्याग्रे श्रीं बीजं कृत्वा तत्र नैवेद्यं संस्थाप्य तुलसीदलं हस्ते गृहीत्वा ॐ चन्द्रमा मनसो जातश्चक्षो सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत। ॐ ॐ नमो नारायणाय। ॐ निर्विषीकरणार्थं तारक्ष्यमुद्रा अमृतीकरणार्थं धेनुमुद्रा पवित्रीकरणार्थं शङ्खमुद्रा ॐ दिग्बन्धनार्थं गदामुद्रां संरक्षणार्थं चक्रमुद्रामिति पञ्चमुद्राः प्रदर्श्यो। ॐ ॐ नमो नारायणाय। ॐ अमृतोपस्तरणमसि स्वाहा। ॐ प्राणात्मने नारायणाय स्वाहा। ॐ अपानात्मने श्रीवासुदेवाय स्वाहा। ॐ व्यानात्मने सङ्कर्षणाय स्वाहा। ॐ उदानात्मने प्रद्युम्नाय स्वाहा। ॐ समानात्मने श्री अनिरुद्धाय स्वाहा। अनिरुद्धाय इदं मम स्वस्य देवस्य च मध्ये वस्त्रं धृत्वा ॐ वासुदेवा परिमेय सुधामन् शुद्ध सदोदित सुंदरीकांत धराधरण धारण वेधुर धर्तः सौधृति दिधृति ते ध्रुविधातः। नैवेद्यं समर्पयामि। नैवेद्यमध्ये पानीयम् उत्तरापोषणं हस्तप्रक्षालनं मुखप्रक्षालनं करोद्वर्तनार्थे चन्दनं मुखवासार्थे पूगीफलताम्बूलं नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिश श्रोत्रात् तथा लोकामकल्पयन् ताम्बूलं समर्पयामि। हिरण्यगर्भगर्भस्थं हेमबीजं विभावसोः अनन्तपुण्यफलदमतः शान्तिं प्रयच्छ मे। हिरण्यपुष्पदक्षिणां समर्पयामि। ॐ सप्तास्यासन् परिधयस्त्रिसप्त समिधः कृताः देवा इति यज्ञं तन्वाना अबध्नन् पुरुषं पशुम्। ॐ मङ्गलं भगवान् विष्णुर्मङ्गलं मधुसूदनः मङ्गलं देवकी पुत्रो मङ्गलं गरुडध्वजः कोटयो ब्रह्महत्यानामगम्यागम्य कोटयः दहत्या लोकमात्रेण विष्णोस्सारार्तिकं मुखम्। ॐ नमो महद्भ्यो नमो अर्भकेभ्यो नमो युवभ्यो नमः यजाम देवान्यदेशक्रमाममाज्याय शस्यं समावृक्ष्य देवाः। ॐ ममत्तु नः परिज्मावतरः ममत्वातो अपामृषिण्णवान् शिशीतमिन्द्रा पर्वतायुवन्नस्तन्नो विश्वे वरिवस्यन्तु देवाः। आरती सकल दवरनो पवित्र काण आरती घेया, तदनंतर हात धुवून पवित्र घाण घेया। ओम ममत्तु न प्रजिमावतरः ममत्वातोपामृषिण्णवान् शिशीतमिन्द्रा पर्वतायुवन्नस्तन्नो विश्वे वरिवस्यन्तु देवाः। कथा ते अग्ने शुचयन्त आयुर्ददाजुर्वाजे प्राणाः उभे यत्तोकेतनयैरदानामृतस्य धामिन्द्रणयन्त देवाः। ॐ यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। म्हणा विद्या बुद्धि धनैश्वर्य पुत्र पौत्रादि संपदः पुष्पांजलि प्रदानेन देहि मे ईप्सितं वरम्। आवाहित महाविष्णवे नमः। मंत्रपुष्पांजलिं समर्पयामि। हे ठिकाणी येऊन प्रदक्षिण काढ नमस्कार करा, राबीलकडे नाही। ओम यानि कानि च पापानि जन्मान्तर्कृतानि च तानि तानि विनश्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसंभवः त्राहि मां कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष मां पुरुषोत्तम। प्रदक्षिण नमस्कारान् समर्पयामि। छत्रादि सर्वे राजोपचारार्थे तुलसीदलं समर्पयामि। हस्ते पुष्पाक्षतान् गृहीत्वा हातांतु तुळसी फूल अक्षत दोर घेऊन देवा येत्रा पाय पडराबा। म्हणा गतं पापं गतं दुःखं गतं दारिद्र्यं एव च आगताः सुख संपत्तिः पुण्योऽहं तव दर्शनात् अपराध सहस्राणि क्रियन्ते अहर्निशं मया तानि सर्वाणि मे देव क्षमस्व पुरुषोत्तम क्षमस्व पुरुषोत्तम क्षमस्व पुरुषोत्तम। प्रार्थनां समर्पयामि। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय इति समर्पयेत अनेन मया मणा संकल्पित लघुविष्णु यज्ञांग आवाहित महाविष्णु प्रीत्यर्थं कृत प्रसन्न पूजनेन भगवान श्री मुख्यप्राण अंतर्गत महाविष्णुः प्रीयतां प्रीतो भवतु। तत्सत् श्री कृष्णार्पणमस्तु। कलशाचेर दवरा कृष्णार्पण म्हणा। प्रमादात् कुर्वतां कर्म प्रत्यवेताध्वरेषु यतः स्मरणादेव तद्विष्णोः सम्पूर्णं स्यादिति श्रुतिः। विष्णवे नमः, विष्णवे नमः, विष्णवे नमः। थंय यज्ञकुंड आहे द्रावच्या। श्री विष्णु प्रेरणया श्रुत प्रीत्यर्थं मया म्हणा संकल्पित लघु विष्णु विधानांग होमं कर्तुं स्थंडिलोल्लेखनाद्यग्नि प्रतिष्ठापनं विहित हवनाख्यं कर्म करिष्ये। गोमयादिलिप्ते शुद्ध देशे शुद्ध मृदा ऐशान्यारंभं उदक संस्थं चतुरस्रं चतुरंगुलोन्नतम् अंगुलोन्नतं वा चतुर्दिक्षु मिलित्वा द्विसप्तत्यंगुलपरिधिकं फलितम् अष्टादशांगुलविस्तृतं होमानुसारेण तदधिकं वा न तु ततो न्यूनं मध्योन्नतं स्थंडिलं कुर्यात्। तद्गोमयेन प्रदक्षिणमुपलिप्य दक्षिणे अष्टौ उदीच्यान्वे प्रतीच्याञ्चतुः प्राच्यामर्धम् इत्यांगुलानि त्यक्त्वा दक्षिणोपक्रमामुदक संस्थां प्रादेशमात्राम् एकां लेखां लिखित्वा तस्याः दक्षिणोत्तरयो प्रागायते पूर्वरेखया असंसृष्टे प्रादेशसंमिते द्वे लेखे लिखित्वा तयोर्मध्ये परस्परसंदृष्टा उदक संस्था प्रागायताः प्रादेशसंमिताः यज्ञीय शकलमूलेन दक्षिणहस्तेनोल्लिख्य रेखासु तच्छकलमुदकग्रन्थिदाय स्थण्डिलम् अद्भिरभ्युक्ष्य आग्नेयान्निरस्य पाणिं प्रक्षाल्य वाग्यतो भवेत्। ओम ब्रह्मज्ञानं प्रथमं प्रोत्साविधीमतस्सुरुचुवेन आवह सबुध्न्या उपमास्य विष्टा सतस्य योनिमसतस्य विवाह। ओम भूर्भुवस्वा ब्रह्मणे नमः। ओम यमाय सोमं सुनयमाय जुहुता हविः यमं ह यज्ञो गच्छत्यग्निरूतो अलङ्कृतः। ओम भूर्भुवस्वा यमाय नमः यमं मावाहयामि। ओम सोमो धेनुं सोमो अर्वन्तमाशुं सोमो वीरं कर्मण्यं ददाति साधन्यं विदथ्यं सभयं पितृश्रवणयो ददाशरस्मै सोमाय नमः सोमं मावाहयामि। ओम कद्रुद्राय प्रचेतसेमि लुष्टमाय तव्यसे ओचेमशन्तमवृधे। ओम भूर्भुवस्वा रुद्राय नमः रुद्रं मावाहयामि। ओम इदं विष्णुरुचक्रमे त्रेधानि दधे पदं समूढमस्य पांसुरे विष्णवे नमः विष्णुं मावाहयामि। ओम इन्द्रं वो विश्वतस्परि हवामहे जनेभ्यः अस्माकमस्तु केवलः शतक्रतुं मावाहयामि। कुण्डे ओम चतुष्कपरदायुवति सुपेशा घृतप्रतीकावयुनानि वस्ते तस्यां सुपर्णावृषणानिषेधतुर्यत्र देवादधिरे भागधेयम्। कुण्डे ओम भूर्भुवस्वा लक्ष्म्यै नमः लक्ष्मीं मावाहयामि। यो नौ ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। श्रीनारायणाय नमः नारायणं मावाहयामि। ब्रह्मायमश्च सोमश्च रुद्र ईशशतक्रतुः पूजनीया क्रमेणैव रेखाणामधिदेवताः रेखादेवताभ्यो नमः। सकलपूजार्थे गन्धाकृतपुष्पं समर्पयामि। ततः अग्निचेरी हळदी कुमकुम घाला यजमानीन। अनेक यज्ञा वेळा यजमानी तशी ततस्तैजसेना संभवे मृन्मयेन वा पात्रयुग्मेन सम्प्रीकृत्य सुवासिन्या श्रोत्रियागारात् स्वगृहाद् वा समृद्धं निर्धूममग्निमारुतं चण्डिलादाग्नेया निधाय। ओम जुष्टो दमूना आत्रेयो वसुश्रुतोऽग्निसृटुभ एह्यग्ने राहुगणो गौतमोऽग्निसृटुभ अग्न्यावाहने विनियोगः। ओम जुष्टो दमूना अतिथिर्दुरोणयमन्नो यज्ञमुपयाहि विद्वान् विश्वा अग्ने अभियुजो विहत्या शत्रूयतामाभरा भोजनानि एह्यग्न इह होतानि वीदादब्धसुभर एता भवानः अवतान् द्वारोदसि विश्वमिन्वेजामहे सोमनसाय देवान् इत्यक्षतेरावाह्य आच्छादनं दूरीकृत्य समस्तव्यार्तीनां परमेष्टि प्रजापतिर्बृहति। अग्निप्रतिष्ठापने विनियोगः। ॐ भूर्भुवस्वः विष्णुवीर्यात्मक बलवर्धन नामानमग्निं प्रतिष्ठापयामि इत्यग्निं प्रतिष्ठाप्य आनीताग्निपात्रे अक्षतोदकं प्रास्य पात्रद्वयम् एकीकृत्य प्रोक्षितेन्द्राणि निक्षिप्य वेणुधमन्यां प्रबोध्य प्रणूनमिति मन्त्राणां हव्यवाहनो जातवेदाग्निस्तृष्टुप इन्धन प्रक्षेपणे विनियोगः। ॐ प्रणूनं जातवेरसमश्वं विनोत वाजिनम् इदन्नो बर्हिरासदे अस्य प्रजातवेरसो विप्रवीरस्य मेळुकाः महिर्मियर्मिसुष्टुतिं यारुचो जातवेरसो देवत्राह व्यवाहनीः ताभिर्नो यज्ञमिन्वतो। ॐ अग्निनाग्निः समिध्यते कविर्गृहपतिर्युवा हव्यवाड्युहास्यः। ॐ अग्निः सप्तिं वाजं भरं ददात्यग्निर्वीरं श्रुत्यं कर्मनिष्ठाम् अग्निरोदसी विचरत्समञ्जन् अग्निर्नारीं वीरकुक्षिं पुरन्धिम् अग्नेरप्नस समिधस्तु भद्रा अग्निर्महीरोदसी आविवेका अग्निरेकञ्चोदयत्समत्स्वग्निर्वृत्राणि दयते पुरोणि अग्निर्हत्यञ्जरतः कर्णमावाग्निरद्भ्यो निरदहज्जरोथम् अग्निरत्र्यङ्घर्म ऊरुह्यदन्तरग्निन्द्रमेदं प्रजया सजसम् अग्निर्दाद्रवीणं वीरपेक्षाग्निर्षिंह्यसहस्रातनोति अग्निर्दिव्यहव्यमाततानाग्निर्धामानि विभृता पुरुत्रा अग्निमुक्थैर्षयो विभयन्ते अग्निर्नरो याम निबाधिता अग्निं वयो अंतरिक्ष पदे पतन्तो अग्निसहस्रा परियाति गोनाम् अग्निं विष ईळते मानुषीर्या अग्निं मनुषो नहुषो विजाताः अग्निर्गान्धर्वीं पथ्यामृतस्याग्निर्गव्यूतिर्घृतानुगता अग्नये ब्रह्मर्भवत तक्षुरग्निर्महामवोचामासु वृत्तिम् अग्ने प्रावजरितारयं विष्टाग्ने महिद्रवीणमायोजस्वा चत्वारि शृङ्गा गौतमो वामदेवो अग्निसृष्टुप अग्निमूर्ति ध्याने विनियोगः। यजमान पायं पडा। ॐ चत्वारि शृङ्गात्रयोऽस्य पादा द्वे शीर्षे सप्तहस्तासोऽस्य त्रिधा बद्धो वृषभोरोर्वेति महोदेवो मर्त्यामाविवेच सप्तहस्तश्चतुशृङ्ग सप्तदिवो द्विशीर्षकः त्रिपात् प्रसन्नवदनः सुखासीन शुचिस्मितः स्वाहान्तु दक्षिणे पार्श्वे देवीं वामे स्वधां तथा बिभ्रद्दक्षिणहस्तैस्तु शक्तिमन्नं सुजन्त्वं तोमरं व्यजनं वामे घृतपात्रं च धारयन् मेषारूढो जटाबद्धो गौरवर्णो महोजतः धूम्रध्वजो लोहिताकः सप्तार्जिः सर्वकामदः आत्माभिमुखमासीन एवं रूपो हुताशनः एष हि देव प्रदिशो नु सर्वाः पूर्वो हि जातः सौगर्भयन्तः सविजायमानः सजनिष्यमाणः प्रत्यङ्मुखा तिष्ठतु विश्वतो मुखः अग्ने वैश्वान्द्र शाण्डिल्यगुरुतरमेघारूढ कपिलजट प्रामुखो देव मम सन्मुखो भव व्याप्तो भव वरदो भव। कुंडाच्या आठ ठिकाण भटमामान सांगितलं तशी अक्षत घाला। ॐ पूर्वे इंद्राय नमः, ॐ अग्नये नमः, ॐ यमाय नमः, ॐ निर्ऋतये नमः, ॐ वरुणाय नमः, ॐ वायवे नमः, ॐ सोमाय नमः, ॐ ईशानाय नमः, मध्ये श्रीयज्ञपुरुषाय नमः। अर्चन्तः हवामहे अर्चन्तः समिधीमहे अग्ने अर्चन्तु हुतये आयान्तु देवं पुरुषं महान्तं सुरासुरैर्ब्रह्महरिश्च रुद्रं देवादयो यज्ञमुखाश्च सर्वे प्रविष्टकुण्डे सुरलोकनाथ अग्नये नमः। सकल पूजार्थे गन्धाक्षतपुष्पं समर्पयामि। क्रियमाणे होमे देवता परिग्रहार्थम् अन्वाधानमहं करिष्ये। समिद्वयमादाय अस्मिन्नन्वाहिते अग्नौ अस्याग्ने यजमानान् आचार्यान् समिध धोरून घेवचे अन्वाधाना समिधा आचार्यान् धोरून घेवचे। ॐ अस्मिन्नन्वाहिते अग्नौ अस्याग्नेः गर्भाधानादि षोडश संस्कार सिद्ध्यर्थं समस्तव्यार्तीनां षोडशवारमाज्येन यक्ष्ये अग्नैर्वैष्णवत्वसिद्ध्यर्थम् अष्टाक्षरमूलमन्त्रेण अष्टवारं विष्णुषडक्षरमन्त्रेण अष्टवारं वासुदेवद्वारशाक्रमन्त्रेण अष्टवारं पुरुषसूक्तेन षोडशऋग्भिः प्रतिऋचा एकैकसङ्ख्यया आज्येन यक्ष्ये जातवेदसमग्निमिद्भेन प्रजापतिं प्रजापतिं चाघारदेवते आज्येन अग्ने सोमो चक्षुषी आज्येन अत्र प्रधानं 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 श्रीलक्ष्मीनृसिंहं नृसिंह प्रधानं गणपतिं गणानात्वेन्ति मन्त्रेण वराहुत्या यक्ष्ये लक्ष्मीनृसिंहं नृसिंहारुटुं मन्त्रेण 32 संख्यया केवल आद्यद्रव्येण यक्ष्ये पुनरत्र प्रधानं प्रधानं श्रीमहाविष्णुम् इदं विष्णुरिति मन्त्रेण 28 वारं तथा च नारायणाष्टाक्षरमूलमन्त्रेण 108 केवल आद्यद्रव्येण यक्ष्ये पुनः संकल्पितलघुविष्णुविधानाङ्गत्वेन नवममण्डलान्तर्गत पवमानस्य 10 शतर्चानां प्रतिरचं तिसृभिः आहुतिभिः घृताक्ततिलद्रव्येण तत्पूर्वं प्रणव व्याहृति गायत्री द्वादशाक्षर पुरुषसूक्तेन च प्रतिमन्त्रम् एकैकसङ्ख्यया घृताक्ततिलद्रव्येण यक्ष्ये पुनः अष्टाक्षरमूलमन्त्रेण 28 संख्यया केवल आद्यद्रव्येण यक्ष्ये विष्णुपीठावरणदेवताः ब्रह्मादि सर्वतो भद्रमण्डलदेवतानाम् एकैकसङ्ख्यया केवल आद्यद्रव्येण यक्ष्ये कर्म मध्ये सम्भावित सकलदोषनिवृत्त्यर्थं न्यूनातिरिक्तदोषप्रायश्चित्तार्थं समस्तव्यार्तिमन्त्रेण 108 संख्यया घृताक्ततिलद्रव्येण यक्ष्ये शेषेण सृष्टकृतम् अग्निमिदमसन्नहनेरुद्रमया समग्निं देवान् विष्णुम् अग्निं वायुं सूर्यं प्रजापतिं च एताः प्रायश्चित्तदेवता आज्येन ज्ञाता ज्ञातदोषनिबर्हणार्थं त्रिवारमग्निमृतश्चाज्येन विश्वान् देवान् संस्रावेण यक्ष्ये अङ्गदेवताः प्रधानदेवताः सर्वाः सन्निहिताः सन्तो एवं साङ्गोपाङ्गेन कर्मणा सद्यो यक्ष्ये समस्तव्यार्तीनां परमेष्ठि प्रजापतिर्बृहति अन्वाधानसमिद्धो मे विनियोगः ॐ भूर्भुवस्व स्वाहा। प्रजापते श्रीवासुदेवाय इदन्न मम अग्न्यायतना दृष्टाङ्गुलपरिमिते देशे ऐशानीं दिशमारभ्य प्रदक्षिणं समन्तात् सोदकेन बाणिना त्रिः परिमृज्य दशाङ्गुलमिते देशे प्राच्यादिषु प्रस्तनीयात् तत्र प्राच्यां प्रतीच्याम् उदगग्राद्रभाः अवाच्यामुदीच्यां च प्रागग्राः पूर्वपश्चात् परिस्तरणमूलयोरुपरि दक्षिणपरिस्तरणम् उत्तरपरिस्तरणं तदग्रयोरधस्तात् अनियत संख्या एकैकस्यां दिशि चत्वारश्चत्वारः इत्येवं 16 वा ततोऽग्नेर्दक्षिणतो ब्रह्मासनार्थम् उत्तरतश्च पात्रासाधनार्थं कांश्चित् प्रागग्रान् दर्भानास्तनीयात् अग्नेः ऐशानतस्त्रिरम्भसा परिषिच्य उत्तरास्तीर्णेषु दर्भेषु तिलस्थाली प्रोक्षिण्यौ दर्वी स्रुवौ प्रणीता आद्यपात्रे इदमा बर्हिषि च इत्येतावतामेव आसादनं ततः प्रोक्षिणीपात्रमुत्तानं कृत्वा तत्रानन्तर्गर्भितसाग्र समस्थूल प्रादेशमात्र कुशद्वय रूपे पवित्रे निधाय शुद्धाभिरद्भिस्तत्पात्रं पूरयित्वा गंधपत्र पुष्प अक्षतान् क्षिप्त्वा हस्तयोरङ्गुष्ठुपृष्टिकाभ्याम् पाणिभ्याम् उदगग्रे पृथक् पवित्रे धृत्वा अपहात्रिरुत्पूय पात्राणि उत्तानानि कृत्वा इध्मञ्च विसृष्य सर्वाणि पात्राणि त्रिप्रोक्षयेत्। ता आपः किञ्चित् कमण्डलौ क्षिपेदित्येके प्रणीता पात्रम् अग्नेः प्रत्यङ्निधाय तत्र प्रागग्रे पवित्रे निधाय शुद्धाभिरद्भिस्तत्पात्रं पूरयित्वा गन्धपत्र पुष्प अक्षतान् निक्षिप्य ब्रह्मन् अपः प्रणेष्यामि इति पृच्छेत्। ॐ बृहस्पतिर्ब्रह्मा ब्रह्म सदन आशिष्यते बृहस्पते यज्ञं गोपाय स यज्ञं गोपाय स यज्ञपतिं पाहि स यज्ञं पाहि स यज्ञपतिं पाहि समां पाहि सदा यज्ञमना एव वर्तेत। ॐ भूर्भुवस्वः बृहस्पति प्रसूतः। ॐ प्रणय इत्यनुजानीयात् कर्ता पूर्णपात्रमुखसममुद्धृत्य अग्नेरुत्तरतो दर्भेषु निधाय ते पवित्रे गृहीत्वा अन्यैर्दर्भैराच्छादयेत्। ततस्ते पवित्रे आज्यपात्रे निधाय तत्पात्रं पुरतः संस्थाप्य तस्मिन्नाज्यमासिच्य अग्नेरुत्तरतस्थिताङ्गारान् भस्मना सहाग्नेः उदक्परिसरणात् बहिर्निरुह्य तेषु आज्यपात्रम् अधिश्रित्य ज्वलता दर्भोन्मुखेनावज्वल्य अङ्गुष्ठपर्वमातरं प्रक्षालितं दर्भाग्रद्वयम्। आज्ये प्रक्षिप्य पुनर्ज्वलता तेनैव दर्भोन्मुखेन हविर्द्रव्यैः सहाज्यं त्रिः पर्यग्निं कृत्वा तदुन्मुखम् अपास्य अपत्पृष्ट्वा आज्यस्थालीं भुवि कर्षयित्वा उदगुद्वास्य अङ्गारान् प्रत्यूह्य अपत्पृष्ट्वा तत्रस्थमेवाज्यं सवितृष्ट्वा हिरण्यस्तूपसविता पुरौष्णिक आज्यस्य उत्पवने नियोगः। ॐ सवितुष्ट्वा प्रसव उत्पुनां यच्छिद्रेण पवित्रेण वसोः सूर्यस्य रश्मिभिः एकवारं द्विस्तूष्णीं प्रोक्ष्य स्वाहा स्कन्दाय इदन्न मम अथाग्ने पश्चात् परिस्तरणात् बहिरात्मनो कृतो भूमिं प्रोक्ष्य तत्र बर्हिः सन्नहनीं रज्जुमुदकक्रां प्रसार्य तस्यां बर्हिः प्रागगरमुदकपवर्गम् अविरलमास्तीर्य तस्मिन् आद्यपात्रं निधाय स्रुवादिसम्मार्जयेत दक्षिणेन हस्तेन सृक्स्रुवौ गृहीत्वा सव्येन कांश्चित् दर्भानादाय सहैवाग्नौ प्रदाप्य सृचन्निधाय स्रुवं वामहस्ते गृहीत्वा दक्षिणहस्तेन स्रुवस्य विलं दर्भाग्रैः प्रादक्षिण्येन प्रागादिप्रागपवर्गं त्रिस्संवृज्य ततो दर्भाणां मूलैः दण्डस्याधस्ताद्बिलपृष्ठादारभ्य यावदुपरिष्टाद्बिलं तावत् त्रिस्संवृज्य अधिभिप्रोक्ष्य स्रुवन्निष्टप्य आद्यादुत्तरतो निधाय जुहुञ्चैवमेव संवृज्य प्रोक्ष्य प्रताप्य स्रुवादुत्तरतो निधाय दर्भान् अद्भिः क्षालयित्वा अग्नावनुप्रहरेत्। ॐ विश्वानिनो दुर्गः जातवेदः सिन्धुन्न नामादूरिताति पर्षे अग्नेयत्रिवन्नमसा गृणानः अस्माकं बोध्यविता तनूनां यस्त्वार्हदा कीर्णामन्यमानः अमर्त्यं मर्त्यो जोह वै मे जातवेदो यशोऽस्मासुधीः प्रजाभिरग्निमृतत्वमश्यां यस्मै त्वं सुकृते जातवेदौ लोकमग्ने कृणवस्योनम् अश्विनं सपुत्रिणं वीरवन्तं गोमन्तं रयिन्न अशते स्वस्ति। अग्नये नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पं समर्पयामि। समस्तव्यार्थीनां परमेष्टि प्रजापतिर्बृहति अग्नेः षोडश संस्कार होमे विनियोगः। ॐ भूर्भुवः स्वः स्वाहा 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 ॐ भूर्भुवः स्वः स्वाहा। प्रजापते श्री वासुदेवाय इदन्न मम। ॐ ॐ नमो नारायणाय स्वाहा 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 ॐ ॐ नमो नारायणाय स्वाहा। श्रीनारायणाय इदन्न मम। ॐ ॐ विष्णवे नमः स्वाहा ॐ विं विष्णवे नमः स्वाहा ॐ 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 विष्णवे नमः स्वाहा। विष्णव इदन्न मम। ॐ ॐ नमो भगवते वासुदेवाय स्वाहा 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 ॐ ॐ नमो भगवते वासुदेवाय स्वाहा। श्री वासुदेवाय इदन्न मम। ॐ सहस्रशीर्षा पुरुष सहस्राकृतसहस्रपात् स भूमिं विश्वतो वृत्वात्यतिष्ठद्दशाङ्गुलं स्वाहा। ॐ पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानो यदन्नेनातिरोहति स्वाहा। ॐ एतावानस्य महिमा तोज्यायांश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि स्वाहा। ॐ त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येह भवत् पुनः ततो विश्वं व्यक्रामत्साशनानशने अभि स्वाहा। ॐ तस्माद् जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमधो पुरस्वाहा। ॐ यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इदमः शरद्धवि स्वाहा। ॐ तं यज्ञं बर्हिषि प्रोक्षन् प्रोषन् जातमकृतः तेन देवा अयजन्तः साध्यार्षयश्च ये स्वाहा। ॐ तस्माद् यज्ञात् सर्वहुतसम्भृतं बृहदाज्यं पशून्तांश्च क्रेवायुव्यानारण्यान् ग्राम्याश्च ये स्वाहा। ॐ तस्माद् यज्ञात् सर्व बहुत सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् यजुस्तस्मात् जायत स्वाहा। ॐ तस्मादश्वाय जायन्त एके चो भयादतः गावोह जज्ञिरे तस्मात् तस्मात् जाता अजावय स्वाहा। ॐ यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्म शरद्धवि स्वाहा। ॐ यत्पुरुषं व्यदधुकृधाव्यकल्पयन्मुखं किमस्य को बाहुका ऊरुपादा उच्येते स्वाहा। ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य वैश्यः पद्भ्यां शूद्रो अजायत स्वाहा। ॐ चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत स्वाहा। ॐ नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकावकल्पयन् स्वाहा। ॐ सप्तास्यासन् परिधयस्त्रिसप्त समितः कृताः देवाय यज्ञं तन्वाना अबध्नन् पुरुषं पशुं स्वाहा। ॐ यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्या सन्ति देवा स्वाहा। परमात्मने इदं न मम अग्नेः परिसमूहनं पर्युक्षणम्। ॐ पीठपूजां करिष्ये। हस्ते तुलसी पुष्पं हस्ते गृहीत्वा मूलपीठमध्ये ॐ ॐ नमो नारायणाय ॐ ॐ पं परदेवतायै नमः ॐ पं परम ॐ ॐ गुङ्गुरुभ्यो नमः ॐ सं सर्वदेवताभ्यो नमः ॐ सं सर्वगुरुभ्यो नमः। आग्नेयादिकोणेषु ॐ गङ्गुरुडाय नमः वेदव्यासाय नमः दुन्दुर्गायै नमः ॐ सं सरस्वत्यै नमः। पादोर्धभागे तेष्वेव कोणेषु धर्माधिपतये ॐ ययमाय नमः ज्ञानाधिपतये वां वायवे नमः वैराग्याधिपतये शिं शिवाय नमः ऐश्वर्या अधिपतये इन्द्राय नमः। पूर्वारितिकुबलकेषु ॐ अधर्माधिपतये निन्निरतये नमः ॐ अज्ञानाधिपतये दुन्दुर्गायै नमः ॐ अवैराग्याधिपतये काङ्कामाय नमः अनैश्वर्याधिपतये रुद्राय नमः। पीठादो मध्यभागे ॐ पं परमपुरुषाय नमः आधाररूपिण्यै शंशक्त्यै नमः ॐ वां वायुकूर्माय नमः ॐ अं अनन्ताय नमः ॐ ब्रह्म पृथिव्यै नमः ॐ क्षीं क्षीरसागराय नमः ॐ श्वें श्वेतद्वीपाय नमः ॐ दिव्यरत्नात्मकमहामण्डपाय नमः मध्ये पं पद्माय नमः षट्कोणमद्मं ध्यात्वा सूर्यमण्डले नारायणाय नमः सोममण्डले विष्णवे नमः हुताशनमण्डले नान्नारसिंहाय नमः देवस्य सव्ये संसत्त्वाभिमानिन्यै श्रीं श्रियै नमः रजोभिमानिन्यै भूं भूम्यै नमः तमोभिमानिन्यै दुन्दुर्गायै नमः पूर्वारिकसोपानेषु ओमात्मने नमः ॐ मम मन्त्रात्मने नमः पं परमात्मने नमः ॐ ज्ञां ज्ञानात्मने नमः ॐ विमलायै नमः ॐ ॐ उत्कर्षण्यै नमः ॐ ज्ञां ज्ञानायै नमः ॐ क्रीं क्रियायै नमः ॐ यों योगायै नमः ॐ प्रं प्रभुयै नमः ॐ संसत्यायै नमः ॐ ईं ईशानायै नमः ॐ अं अनुग्रहायै नमः योगपीठस्वरूपात्मने अं अनन्ताय नमः विष्णोरासनभूताय दिव्यरत्नमयाय च प्रधानपुरुषेशाय महापीठाय ते नमः। आसनादिकं देवेन सह दद्यात्। ॐ पांपडा अङ्गारवर्णभितोण्डभिप्राभिव्याप्तं परश्वदधनुर्धरमेकवीरं ध्यायेद जय च पुरुहूतो मुखैस्तुवद्भिः आवीतमात्मपदवीं प्रतिपादयन्तं संहर्ता सर्वदोषाणामग्निस्तः सर्वदाहकः नित्यानन्दोऽग्निवर्णश्च रामः परुगवृत्सदा ए हिरविरत्पद्मस्थितः श्रीपुरुषोत्तम आवाहयामि अग्नो त्वां प्रतिमायां रमापते। ॐ आत्मा देवानां भुवनस्य गर्भो यथा वशं च रतिदेव एषः घोषायुधस्य शृण्वीरेण रूपं तस्मै वाताय हविषा विधेम रविहृत् पद्मस्र श्री मुख्य प्राणान्तर्गत परशुराम ए हे आगच्छागच्छ भगवन्तं परशुरामम् अस्मिन्नग्नौ आवाहयामि। ॐ ॐ नमो नारायणाय ॐ आवाहितो भव संस्थापितो भव सन्निहितो भव सन्निरुद्धो भव सन्मुखो भव अवकुण्ठितो भव पूजाङ्ग्रहाण प्रसीद प्रसीद तप्तजाम्बूर्णप्रख्यं शङ्खचक्रगदामुजैः लसच्चतुर्भुजं शान्तं पद्मकिञ्जल्कवासदं स्फुरत्किरीटकटककटिसूत्रवराङ्गदं श्रीवत्सवक्कसम्भ्राजत् कौस्तुभं मनमारिणं परशुरामाय नमः ध्यायामि। ॐ सहस्रशीर्षा पुरुष सहस्राक सहस्रपात् स भूमिं विश्वतो वृत्वात् अतिष्ठद्दशाङ्गुलम्। ॐ पुरुष एवेदं सर्वयद्भूतं यच्च भव्यम् उतामृतत्वस्येषानो यदन्नेनातिरोहति। ॐ एतावानस्य महिमातोऽध्यायांश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि। ॐ त्रिपादूर्ध्वबुधैः पुरुषः पादोऽस्यः भवत् पुनः ततो विश्वं व्यक्रामत्साशनानशने अभि। ॐ तस्माद् विराळ जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः। ॐ यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्या आसीदाज्यं ग्रीष्म इद्मश्रद्धभिः ॐ तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्तः साध्यार्हयश्चये ॐ तस्माद्यज्ञात् सर्वभूतसंभृतं बृहदाज्यं पशून्तांश्चक्रे वायव्यानारण्यान् ग्राम्याश्चये ॐ तस्माद्यज्ञात् सर्वभूतरजः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्यजुस्तस्माद् जायत ॐ तस्मादश्वाय जायन्त एके चोभयादतः गावोह जज्ञिरे तस्मात् तस्मात् जाता अजावयः। स्वाहा स्वधाभ्यां नमः। हरिद्रां कुङ्कुमं समर्पयामि। आवरणपूजां करिष्ये। मध्ये ओम श्री नारायणाय नमः। वामे लक्ष्मीं नमः। दक्षिणे धन्धराय नमः। प्रथमावरणं समर्पयामि। पूर्वार्चतुर्दिक्षो ओम क्रंक्रद्धोलकाय नमः। मम महोलकाय नमः। वीं वीरोलकाय नमः। द्युन्द्युलकाय नमः। आग्नेयादिकोणेषु ओम तं सहस्रोलकाय नमः। ओम तं सहस्रोलकाय नमः। ओम तं सहस्रोलकाय नमः। ओम तं सहस्रोलकाय नमः। द्वितीयावरणं समर्पयामि। पूर्वार्चतुर्दिक्षो ओम क्रंक्रद्धोल ओम वाम वासुदेवाय नमः। सं संकृष्णाय नमः। ओम ब्रह्म प्रद्युम्नाय नमः। ओम अनिरुद्धाय नमः। आग्नेयादिकोणेषु मां मायायै नमः। ओम जञ्जयाय नमः। ओम कृङ्कृत्यै नमः। ओम शां शान्त्यै नमः। तृतीयावरणं समर्पयामि। पूर्वार्चतुर्दिक्षो द्वौ द्वौ कोणेषु चैकैकम् ओम कें केशवाय नमः। ओम नारायणाय नमः। ओम मां माधवाय नमः। गोविन्दाय नमः। ओम विष्णवे नमः। मम मधुसूदनाय नमः। ओम चन्द्रविक्रमाय नमः। ओम वाम वामनाय नमः। ओम श्रीं श्रीधराय नमः। ओम रं ऋषिकेशाय नमः। ओम पं पद्मनाभाय नमः। ओम दां दामोदराय नमः। चतुर्थावरणपूजां समर्पयामि। पूर्वार्चतुर्दिक्षो द्वौ कोणेषु एकैकम् ओम मम मत्स्याय नमः। ओम कूर्माय नमः। ओम मम राहाय नमः। ओम नान्नारसिंहाय नमः। ओम वाम वामनाय नमः। ओम भां भार्गवाय नमः। ओम राम राघवाय नमः। ओम कृं कृष्णाय नमः। ओम बुं बुद्धाय नमः। ओम कंकल्किने नमः। ओम मम अनन्ताय नमः। ओम विं विश्वरूपाय नमः। पञ्चमावरणपूजां समर्पयामि। ओम पूर्वार्चतुर्दिक्षो ओम अं अनन्ताय नमः। ब्रह्म ब्रह्मणे नमः। ओम वां वायवे नमः। ओम ईं ईशानाय नमः। आग्नेयादिकोणेषु वां वारुण्यै नमः। गां गायत्र्यै नमः। भां भारत्यै नमः। ओम गिङ्गिरिजायै नमः। ओम गङ्गरुडाय नमः। तद्वामपार्श्वे ओम सौं सौपर्ण्यै नमः। षष्ठावरणं समर्पयामि। पूर्वाद्यष्टदिक्षो ओम इम्मिन्द्राय नमः। ओम अं अग्नये नमः। ओम यञ्यमाय नमः। निन्निर्तये नमः। ओम वं वरुणाय नमः। ओम वां वायवे नमः। ओम सोमाय नमः। ओम ईमीशानाय नमः। ओम निरतिवर्णयोर्मध्ये अमनन्ताय नमः। ईशेन्द्रियोर्मध्ये ब्रह्म ब्रह्मणे नमः। सप्तमावरणपूजां समर्पयामि। आवरणदेवताभ्यो नमः। दशोपचारार्थे गन्धाकृतपुष्पं समर्पयामि। ओम यत्पुरुषं विदधुकरिधाव्यकल्पयन् मुखं किमस्य गौ बाहू का ऊरुपादा उच्येते धूपं समर्पयामि। ओम ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य वैश्यः पद्भ्यां शूद्रो अजायत। दीपं समर्पयामि। दीपान्त उपचारपूजनेन भगवान् यज्ञन्तर्गत परशुरामः प्रीयतां तत्सत्श्री कृष्णार्पणमस्तु। अग्निं परिसमूह्य परिषिच्य ओम अट्टदिका नक्षत ओम विश्वानिनो दुर्गः जातवेदः सिन्धुन्नावादुरिताति वर्षे ओम अग्ने अत्र नमसा गृणानः ओम अस्माकं बोध्यवितातनूनाम् ओम यस्वाहृदा किरणामन्यमानः ओम अमर्त्यं मर्त्योजोह विमे ओम जातवेदोषोऽस्मासु देहि ओम प्रजाभिरग्निमृतत्वमश्याम् ओम यस्मै त्वं सुकृते जातवेदौ लोकमग्ने गृणवस्योनम् अश्विनं सपुत्रणं वीरवन्तं गोमन्तं रयिनाशनये स्वस्ति। आत्मानं च अलङ्कृत्य हस्तं प्रक्षाल्य इदमबन्धनरज्जुमिदमस्थाने निधाय पाणिना इदममादाय मूलमध्याग्रेषु स्रुवेण त्रिरभिघार्य मूलमध्ययोर्मध्यभागे गृहीत्वा अयन्ते वामदेवो जातवेदाग्निस्तृष्टुप इदमहवने विनियोगः। आचार्य हस्ते आचार्य अंदरचे ओम अयंत इदम आत्मा जातवेदस्तेनेध्यस्व वर्धस्व चेद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनानाद्येन समेधय स्वाहा। इदमा जातवेदसे अग्नय इदन्न मम वायव्यकोणमारभ्य आग्नेयकोणपर्यन्तं स्वाहा। प्रजापतय इदन्न मम नैरतगुणतैशानि पर्यन्तं स्वाहा। प्रजापतय इदन्न मम उत्तरे अग्नये स्वाहा। अग्नय इदन्न मम दक्षिणे सोमाय स्वाहा। सोमाय इदन्न मम म्हणा इमानि उपकल्पितानि हवनीय द्रव्याणि यायाः यक्ष्यमाण देवताः ताभ्यः ताभ्यः उद्दिश्य आचार्येण अन्वाधान उक्त संख्यया हुतानि होष्यमाणानि मया सकृदेव परित्यक्तानि न मम यथा दैवतम् अस्तु। गणानान्त्वाशं नकोगत्समदो गणपतिर्जगति वराहुति होमे विनियोगः। ॐ गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नूतिभिः सीदसादनं स्वाहा। गणपति अंतर्गत श्री विश्वंभराय इदं न मम। अस्य श्रीन्द्रसिंह दोगलोक अस्य श्रीन्द्रसिंहारुष्टमन्त्रस्य ब्रह्मार्षि अनुष्टुप्छन्दा लक्ष्मीन्द्रसिंहो देवता हवने विनियोगः। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। मणा श्री लक्ष्मी नृसिंहाय इदं न मम। इदं विष्णुः काणो मेधातिथिर्विष्णुर्गायत्री महाविष्णुप्रीत्यर्थं हवने विनियोगः। ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पांसुरे स्वाहा। दुगिलोक ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पांसुरे स्वाहा। ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पांसुरे स्वाहा। ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पांसुरे स्वाहा। ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पांसुरे स्वाहा। ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पांसुरे स्वाहा। ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पांसुरे स्वाहा। समूढमस्य पांसुरे स्वाहा। विष्णव इदं न मम। दोगे। ॐ अस्य श्रीनारायणाष्टाक्षरमन्त्रस्य अन्तर्यामि ऋषि देवी गायत्रीन्दादि लक्ष्मीनारायणो देवता श्रीमहाविष्णुप्रीत्यर्थं हवने विनियोगः। ॐ ॐ नमो नारायणाय स्वाहा। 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 ओम ओम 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 नमो नारायणाय स्वाहा। स्वाहा श्री नारायणाय इदं मम। हांगा मागशी आतां उपहार घेवचे वचचे भटमामान हांगा यज्ञ मंटपा मागशी 10 मिनिट टायम उठाया पवित्र काणो भटमामाले दिया यजमान उठाया तशी परत 10 मिनिटान हांगा येवन बसचें पवमानाची होम सुरू जाता। तुका म्हणे नाम तुका म्हणे तुका म्हणे नाम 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 तुका म्हणे नाम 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 राम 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 तुका म्हणे नाम तुका म्हणे नाम चैतन्य हे निज धाम चैतन्य हे निज धाम चैतन्य हे निज धाम चैतन्य हे निज धाम नाम घेता न लगे मोल नाम घेता न लगे मोल नाम घेता न लगे मोल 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 नाम घेता न लगे मोल नाम मंत्र नाही खोल नाम मंत्र नाही खोल नाम मंत्र नाही खोल नाम घेता न लगे मोल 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 न लगे मोल न लगे मोल जय राम जय राम जय जय राम श्री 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 राम जय राम जय जय राम राम श्री राम जय राम श्री राम राम जय राम जय जय राम श्री राम जय राम जय जय राम। ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು, ಈ ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು, ಈ ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು, ಈ ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು. ಈ ಕಾಗದವನ್ನು ಓದಿಕೊಂಡು ಕಾಲ ಕಳೆಯಿರೋ, ಈ ಕಾಗದವನ್ನು ಓದಿಕೊಂಡು ಕಾಲ ಕಳೆಯಿರೋ. ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು, ಈ ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು. ಹರೇ ರಾಮ ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ, ಹರೇ ರಾಮ ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ. ಬಿಡಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಕಾಮಕ್ರೋಧ ಬಿಡಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಹೇ ಅಷ್ಟೇ ಇರಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಕಾಮಕ್ರೋಧ ಬಿಡಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ನೇಮಾನಿಷ್ಟೊಳಿರಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಕಾಮಸ ಜನರ ಕೂಡಿದರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಕಾಮಸ ಜನರ ಕೂಡಿದರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಕಾಮಸ ಜನರ ಕೂಡಿದರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ನಮ್ಮ ಕಾಮನಯ್ಯನು ತಾನೇ ಬರೆದ ಕಾಗದ ಬಂದಿದೆ. ನಮ್ಮ ಕಾಮನಯ್ಯನು ತಾನೇ ಬರೆದ ಕಾಗದ ಬಂದಿದೆ. ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು. ಈ ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು. ಹರೇ ರಾಮ ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ. ಹರೇ ರಾಮ ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ. ಹೆಣ್ಣಿನಾಸೆ ಬಿಡಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಹೊನ್ನಿನಾಸೆ ಬಿಡಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಹೆಣ್ಣಿನಾಸೆ ಬಿಡಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಹೊನ್ನಿನಾಸೆ ಬಿಡಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಹೆಣ್ಣಿನಾಸೆ ಬಿಡಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಹೊನ್ನಿನಾಸೆ ಬಿಡಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಮಣ್ಣಿನಾಸೆ ಬಿಡಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಮಣ್ಣಿನಾಸೆ ಬಿಡಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಮಣ್ಣಿನಾಸೆ ಬಿಡಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ನಮ್ಮ ಕಾಮನಯ್ಯನೋ ತಾನೇ ಬರೆದ ಕಾಗದ ಬಂದಿದೆ. ನಮ್ಮ ಕಾಮನಯ್ಯನೋ ತಾನೇ ಬರೆದ ಕಾಗದ ಬಂದಿದೆ. ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು. ಈ ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು. ಹರೇ ರಾಮ ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ. ಹರೇ ರಾಮ ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ. ಹೆಜ್ಜೆ ಕಾಲ ಕಟ್ಟಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಹೆಜ್ಜೆ ಹೆಜ್ಜೆಗೂ ಹರಿನಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಹೆಜ್ಜೆ ಕಾಲ ಕಟ್ಟಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಹೆಜ್ಜೆ ಹೆಜ್ಜೆಗೂ ಹರಿಯನ್ನಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಹೆಜ್ಜೆ ಕಾಲ ಕಟ್ಟಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಹೆಜ್ಜೆ ಹೆಜ್ಜೆಗೂ ಹರಿನಿರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಲಜ್ಜೆ ಬಿಟ್ಟು ಕುಣೀರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಲಜ್ಜೆ ಬಿಟ್ಟು ಕುಣೀರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ಲಜ್ಜೆ ಬಿಟ್ಟು ಕುಣೀರೆಂಬೋ ಕಾಗದ ಬಂದಿದೆ. ನಮ್ಮ ಪುರಂದರ ವಿಠಲನು ತಾನೇ ಬರೆದ ಕಾಗದ ಬಂದಿದೆ. ನಮ್ಮ ಪುರಂದರ ವಿಠಲನು ತಾನೇ ಬರೆದ ಕಾಗದ ಬಂದಿದೆ. ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು. ಈ ಕಾಗದ ಬಂದಿದೆ ನಮ್ಮ ಕಮಲನಾಭನದು. ಹರೇ ರಾಮ ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ. ಹರೇ ರಾಮ ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ. ಹರೇ ರಾಮ ಹರೇ ಕೃಷ್ಣ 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 ಹರೇ ಹರೇ. ರಾಮ ರಾಮ ಹರೇ ಹರೇ ಕೃಷ್ಣ ಕೃಷ್ಣ ಹರೇ ಹರೇ. जेव्हा चराचर तेव्हा होते पंढरपूर. जेव्हा नवत्या गोदा गंगा जेव्हा नवत्या गोदा गंगा तेव्हा होती चंद्रभागा. चंद्रभागेचे ते तटी चंद्रभागेचे तटी। अविनाशी गोमटे आदी रचिली पंढरे मग वैकुंठ नगरे आदी रचिली पंढरे मग वैकुंठ नगरे आदी हो रचिली पंढरे मग वैकुंठ नगरे। जेव्हा नवत्या चराचर जेव्हा नवत्या चराचर तेव्हा होते पंढरपूर। जेव्हा नवत्या गोदा गंगा जेव्हा नवत्या गोदा गंगा जेव्हा नवत्या गोदा गंगा तेव्हा होती चंद्रभागा तेव्हा होती तेव्हा होती चंद्रभागा चंद्रभागेचे तटी चंद्रभागेचे तटी अविनाशी गोमटे आदी रचिली पंढरे मग वैकुंठ नगरे आदी रचिली पंढरे मग वैकुंठ नगरे। नाम्हा म्हणे बा श्री हरी नाम्हा म्हणे बा श्री हरी नाम्हा म्हणे बा श्री हरी श्री हरी नाम्हा नाम्हा म्हणे नाम्हा म्हणे नाम्हा म्हणे नाम्हा म्हणे बा श्री हरी नाम्हा नाम्हा म्हणे बा श्री हरी नाम्हा म्हणे बा श्री हरी तेव्हा देखिली पंढरी तेव्हा तेव्हा देखिली पंढरी चंद्रभागेचे तटी चंद्रभागेचे तटी अविनाशी गोमटे आदी रचिली पंढरे मग वैकुंठ नगरे आदी रचिली पंढरे मग वैकुंठ नगरे। देव्हा नवत्या चराचर देव्हा नवत्या चराचर तेव्हा होते पंढरपूर तेव्हा होते पंढरपूर। देव्हा नवत्या गोदा गंगा देव्हा नवत्या गोदा देव्हा नवत्या गोदा गंगा तेव्हा होती चंद्रभागा तेव्हा होती चंद्रभागा चंद्रभागेचे तटी अविनाशी गोमटे आदी रचिले पंढरे मग वैकुंठ नगरे आदी रचिले पंढरे मग वैकुंठ नगरे मग वैकुंठ नगरे मग वैकुंठ नगरी। Yeah. ವಿಠೋಬನು ಇರುವುದು ನದಿ ತೀರ, ವಿಠೋಬನು ಇರುವುದು ನದಿ ತೀರ, ಅಲ್ಲಿ ಪಂಢರಿ ಭಜನೆಯೇ ವ್ಯಾಪಾರ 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 ವ್ಯಾಪಾರ. ಪಂಡರಾಪುರವೆಂಬ ದೊಡ್ಡ ನಗರ, ಪಂಡರಾಪುರವೆಂಬ ದೊಡ್ಡ ನಗರ, ಅಲ್ಲಿ ವಿಠೋಬನೆಂಬ ದೊಡ್ಡ ಸಾಹುಕಾರ. ಪಂಡರಾಪುರವೆಂಬ ದೊಡ್ಡ ನಗರ, ಅಲ್ಲಿ ವಿಠೋಬನೆಂಬ ದೊಡ್ಡ ಸಾಹುಕಾರ. ವಿಠೋಬನಿರುವುದು ನದಿ ತೀರ, ವಿಠೋಬನಿರುವುದು ನದಿ ತೀರ, ವಿಠೋಬನು ಇರುವುದು ನದಿ ತೀರ, ವಿಠೋಬನಿರುವುದು ನದಿ ತೀರ. ಅಲ್ಲಿ ಪಂಢಾರಿ, ಅಲ್ಲಿ ಪಂಢಾರಿ, ಅಲ್ಲಿ ಪಂಢಾರಿ ಭಜನೆ ವ್ಯಾಪಾರ. ಪಂಡರಾಪುರವೆಂಬ ದೊಡ್ಡ ನಗರ, ಪಂಡರಾಪುರವೆಂಬ ದೊಡ್ಡ ನಗರ, ಅಲ್ಲಿ ವಿಠೋಬನೆಂಬ ದೊಡ್ಡ ಸಾಹುಕಾರ, ಅಲ್ಲಿ ವಿಠೋಬನೆಂಬ ದೊಡ್ಡ ಸಾಹುಕಾರ. ಜೈ ಜೈ ವಿಠಲ ಪಾಂಡುರಂಗ, ಜಯ ಹರಿ ವಿಠಲ ಪಾಂಡುರಂಗ, ಜೈ ಜೈ ವಿಠಲ ಪಾಂಡುರಂಗ, ಜಯ ಹರಿ ವಿಠಲ ಪಾಂಡುರಂಗ. ತಾಯಿ ನೀನೆ ಪಾಂಡುರಂಗ, ತಂದೆ ನೀನೆ ತಾಯಿ ನೀನೆ ಪಾಂಡುರಂಗ, ನಮ್ಮ ಬಂಧು ನೀನೆ ಬಳಗ ನೀನೆ ಪಾಂಡುರಂಗ, ನಮ್ಮ ಬಂಧು ನೀನೆ ಬಳಗ ನೀನೆ ಪಾಂಡುರಂಗ, ತಂದೆ ನೀನೆ ತಾಯಿ ನೀನೆ ಪಾಂಡುರಂಗ, ತಂದೆ ನೀನೆ ತಾಯಿ ನೀನೆ ಪಾಂಡುರಂಗ, ನಮ್ಮ ಬಂಧು ನೀನೆ ಬಳಗ ನೀನೆ ಪಾಂಡುರಂಗ, ನಮ್ಮ ಬಂಧು ನೀನೆ ಬಳಗ ನೀನೆ ಪಾಂಡುರಂಗ. ಭಕ್ತರ ಪೋಷಕ ಪಾಂಡುರಂಗ, ಭಕ್ತರ ಪೋಷಕ ಪಾಂಡುರಂಗ, ಭಕ್ತರ ಪೋಷಕ ಪಾಂಡುರಂಗ, ನಮ್ಮ ಮುಕ್ತಿದಾಯಕ ಪಾಂಡುರಂಗ. ಪಂಡರಾಪುರವೆಂಬ ದೊಡ್ಡ ನಗರ, ಪಂಡರಾಪುರವೆಂಬ ದೊಡ್ಡ ನಗರ, ಅಲ್ಲಿ ವಿಠೋಬನೆಂಬ ದೊಡ್ಡ ಸಾಹುಕಾರ, ಅಲ್ಲಿ ವಿಠೋಬನೆಂಬ ದೊಡ್ಡ ಸಾಹುಕಾರ. ಜೈ ಜೈ ವಿಠಲ ಪಾಂಡುರಂಗ, ಜೈ ಹರಿ ವಿಠಲ ಪಾಂಡುರಂಗ, ಜೈ ಜೈ ವಿಠಲ ಪಾಂಡುರಂಗ, ಜಯ ಹರಿ ವಿಠಲ ಪಾಂಡುರಂಗ. ವಿಠೋಬನಿಗೆ ಪ್ರಿಯ ತುಳಸಿಹಾರ, ವಿಠೋಬನಿಗೆ ಪ್ರಿಯ ತುಳಸಿಹಾರ, ಅಲ್ಲಿ ಭಕ್ತ ಜನರ ವ್ಯಾಪಾರ, ಅಲ್ಲಿ ಭಕ್ತ ಜನರ ವ್ಯಾಪಾರ. ವಿಠೋಬನಿಗೆ ಪ್ರಿಯ ತುಳಸಿಹಾರ, ವಿಠೋಬನಿಗೆ ಪ್ರಿಯ ತುಳಸಿಹಾರ, ಅಲ್ಲಿ ಭಕ್ತ ಜನರ ವ್ಯಾಪಾರ, ಅಲ್ಲಿ ಭಕ್ತ ಜನರ ವ್ಯಾಪಾರ. ವಿಠೋಬನಿಗೆ ಪ್ರಿಯ ಬುಕ್ಕೆಯ ಗಂಧ, ವಿಠೋಬನಿಗೆ ಪ್ರಿಯ ಬುಕ್ಕೆ, ವಿಠೋಬನಿಗೆ ಪ್ರಿಯ ಬುಕ್ಕೆಯ ಗಂಧ, ಅಲ್ಲಿ ಚಂದ್ರಭಾಗ ಸ್ನಾನ ಬರುವಾನಂದ. ಪಂಡರಾಪುರವೆಂಬ ದೊಡ್ಡ ನಗರ, ಪಂಡರಾಪುರವೆಂಬ ದೊಡ್ಡ ನಗರ, ಅಲ್ಲಿ ವಿಠೋಬನೆಂಬ ದೊಡ್ಡ ಸಾಹುಕಾರ, ಅಲ್ಲಿ ವಿಠೋಬನೆಂಬ ದೊಡ್ಡ ಸಾಹುಕಾರ. ಜೈ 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 ವಿಠಲ ಪಾಂಡುರಂಗ, ಜಯ ಹರಿ ವಿಠಲ ಪಾಂಡುರಂಗ ರಂಗ ರಂಗ, ಜೈ ಜೈ ವಿಠಲ ಪಾಂಡುರಂಗ, ಜೈ ಹರಿ ವಿಠಲ ಪಾಂಡುರಂಗ. ಹರಿ ವಿಠಲ ಪಾಂಡುರಂಗ, ಜಯ ಹರಿ ವಿಠಲ ಪಾಂಡುರಂಗ, ಜಯ ಹರಿ ವಿಠಲ ಪಾಂಡುರಂಗ. सखे चल ग सखे पंढरीला, चल ग सखे चल ग सखे पंढरीला। ತಂದೆ ವಾಸುದೇವನಂತೆ ತಾಯಿ ದೇವಕಿಯಂತೆ, ತಂದೆ ವಾಸುದೇವನಂತೆ ತಾಯಿ ದೇವಕಿಯಂತೆ, ದ್ವಾರಕಾ ನಗರವಂತೆ ಗೋಪಿಕಾ ಸ್ತ್ರೀಯರಂತೆ, ದ್ವಾರಕಾ ನಗರವಂತೆ ಗೋಪಿಕಾ ಸ್ತ್ರೀಯರಂತೆ, ದ್ವಾರಕಾ ನಗರವಂತೆ ಗೋಪಿಕಾ ಸ್ತ್ರೀಯರಂತೆ, ದ್ವಾರಕಾ ನಗರವಂತೆ ಗೋಪಿಕಾ ಸ್ತ್ರೀಯರಂತೆ, ನಳಿನ ನಯನ ಕೃಷ್ಣನಂತೆ ಕೊಲ್ಲರಿವರ ಗೆಳೆಯರಂತೆ, ನಳಿನ ನಯನ ಕೃಷ್ಣನಂತೆ ಕೊಲ್ಲರಿವರ ಗೆಳೆಯರಂತೆ, ಅಣ್ಣ ಬಲರಾಮನಂತೆ ಬೆಣ್ಣೆ ತಿಂದ ಚತುರನಂತೆ, ಅಣ್ಣ ಬಲರಾಮನಂತೆ ಬೆಣ್ಣೆ ತಿಂದ ಚತುರನಂತೆ, ಕೋಲನಾಡುವ ಕೋಲನಾಡುವ ಕೋಲು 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 ಗಂಗ ಕೋಲನಾಡುವ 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 ಕೋಲು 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 ಗಂಗ ಕೋಲನಾಡುವ. ಗೆಜ್ಜೆ ಕಟ್ಟಿ ತಾಳ ಹಿಡಿದು ಭಜನೆ ಮಾಡುವ, ಗೆಜ್ಜೆ ಕಟ್ಟಿ ತಾಳ ಹಿಡಿದು ಭಜನೆ ಮಾಡುವ. ಹರಿ ವಿಠ್ಠಲ್ ಜೈ ವಿಠ್ಠಲ್, ಹರಿ ವಿಠ್ಠಲ್ ಜೈ ವಿಠ್ಠಲ್ ಎಂದು ಕುಣಿಯುವ, ಹರಿ ವಿಠ್ಠಲ್ ಎಂದು ಕುಣಿಯುವ. ಪೂರ ಭಕ್ತರೇ ಸಾಧು ಸಂತರೇ, ಪೂರ ಭಕ್ತರೇ ಸಾಧು ಸಂತರೇ, ನಮ್ಮೂರ ಮನೆ ಮನೆಯ ದೇವ ಭಕ್ತರೇ, ನಮ್ಮೂರ ಮನೆ ಮನೆಯ ದೇವ ಭಕ್ತರೇ, ಕೋಲನಾಡುವ ಕೋಲನಾಡುವ ಕೋಲು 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 ಗಂಗಾ ಕೋಲನಾಡುವ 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 ಕೋಲು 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 ಗಂಗಾ ಕೋಲನಾಡುವ. विठ्ठला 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 दीनाची माऊली आजी म्या डोळा देखियली, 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 कर ठेवून। कटी कर ठेवूनिया कटी कर ठेवूनिया कटी कर ठेवूनिया कटी। उभी राहे विठेवरी उभे राहे विठेवरी उभे राहे विठेवरी उभे राहे विठेवरी उभे राहे विठेवरी उभी राहे विठेवरी उभे राहे विठेवरी उभे राहे विठेवरी उभी राहे विठेवरी दीनाची माऊली आजी म्या डोळा देखियली दीनाची माऊली आजी म्या डोळा देखियली दीनाची माऊली आजी म्या डोळा देखियली। मुकुट रत्नाचा साजिरा मुकुट रत्नाचा मुकुट रत्नाचा साजिरा मुकुट साजिरा साजिरा विठ्ठला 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 मुकुट रत्नाचा साजिरा मुकुट रत्नाचा साजिरा वरी मोतियाचा तुरा वरी मोतियाचा तुरा वरी मोतियाचा तुरा वरी मोतियाचा तुरा रूप लावण्य गोदिरे रूप लावण्य रूप लावण्य गोदिरा हृदय पदक साजिरे हृदय पदक साजिरे पदक साजिरे हृदय पदक साजिरे हृदय पदक साजिरे हृदय पदक साजिरे हृदय पदक साजिरे दीनाची माऊली आजी म्या डोळा देखियली दीनाची माऊली आजी म्या डोळा देखियली दीनाची माऊली आजी म्या डोळा देखियली। कासे पिवळा पीतांबर कासे पिवळा पीतांबर कासे पिवळा पीतांबर कासे पिवळा पीतांबर प म प ग ग म प नी the प the म प सा ग सा नि the प म ग ग ग ग सा आ विठ्ठला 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 विठ्ठल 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 विठ्ठला कासे पिवळा पीतांबर कासे पिवळा पीतांबर चरणी त्रिदाचा तोडर चरणी चरणी त्रिदाचा तोडर चरणी त्रिदाचा तोडर भक्ता कृपेची सावली नामावंदी पाय धुळी भक्ता कृपेची सावली नामावंदी भक्ता कृपेची सावली नामावंदी पाय धुळी भक्ता कृपेची सावली नामावंदी पाय धुळी दीनाची माऊली आजी म्या डोळा देखियली दीनाची माऊली आजी म्या डोळा देखियली। दिनाची माऊली आजिना डोळा देखियली कर ठेवूनिया कटी कर ठेवूनिया कटी कर उभी राहे विठेवरी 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 उभे राहे विठेवरी उभे राहे विठेवरी दिनाची माऊली आजिन्या डोळा देखियली दिनाची माऊली विठ्ठला विठ्ठला माया बापा विठ्ठला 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 विठ्ठला। नामदेव कीर्तन करी प्रेम भरे नाचे पांडुरंग। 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 जनाबाही म्हणे देवा बोले अभंग। जनाबाई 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 म्हणे देवा बोले अभंग। नामदेव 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 कीर्तन करी प्रेम भरे नाचे पांडुरंग। नामदेव कीर्तन करी प्रेम भरे नाचे पांडुरंग। अभंग बोलता कीर्तनी रंग ओढवला। अभंग बोलता कीर्तनी रंग ओढवला। अभंग बोलता कीर्तनी रंग ओढवला। प्रेमाचिया चंगे देवा नाचू लागला। प्रेमाचिया चंगे देवा नाचू लागला। प्रेमाचिया चंगे देवा नाचू लागला। नामदेव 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 कीर्तन करी प्रेम भरे नाचे पांडुरंग। नामदेव कीर्तन करी प्रेम भरे नाचे पांडुरंग। नाचत डोलत देवाच्या कळल पीतांबर। नाचत डोलत। पांडुरंग विठ्ठल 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 पांडुरंग। ಹರಿನಾಮ ಜಿಹ್ವೆಯೊಳಿರಬೇಕು ನರನಾದ ಮೇಲೆ ಹರಿನಾಮ ಜಿಹ್ವೆಯೊಳಿರಬೇಕು ನರನಾದ ಮೇಲೆ ಹರಿನಾಮ ಜಿಹ್ವೆಯೊಳಿರಬೇಕು ನರನಾದ ಮೇಲೆ ಹರಿನಾಮ ಜಿಹ್ವೆಯೊಳಿರಬೇಕು ನರನಾದ ಮೇಲೆ ಹರಿನಾಮ ಜಿಹ್ವೆಯೊಳಿರಬೇಕು. ಭೂತದ ಯಾಪರನಾಗಿರಬೇಕು ಪಾತಕವೆಲ್ಲ ಕಳೆಯಲು ಬೇಕು ಭೂತದ ಯಾಪರನಾಗಿರಬೇಕು ಭೂತದ ಯಾಪರನಾಗಿರಬೇಕು ಪಾತಕವೆಲ್ಲ ಕಳೆಯಲು ಬೇಕು ಮಾತು ಮಾತಿಗೆ ಹರಿಯನಬೇಕು ಮಾತು ಮಾತಿಗೆ ಹರಿಯನಬೇಕು ಮಾತು ಮಾತಿಗೆ ಹರಿಯನಬೇಕು ನರನಾದ ಮೇಲೆ ಹರಿನಾಮ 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 ಜಿಹ್ವೆಯೊಳಿರಬೇಕು ನರನಾದ ಮೇಲೆ ಹರಿನಾಮ ಜಿಹ್ವೆಯೊಳಿರಬೇಕು ನರನಾದ ಮೇಲೆ ವೇದಶಾಸ್ತ್ರವನ್ನೋದಲು ಬೇಕು ಭೇದಾಭೇದವ ತಿಳಿಯಲು ಬೇಕು ವೇದಶಾಸ್ತ್ರವನ್ನೋದಲು ಬೇಕು ಭೇದಾಭೇದವ ತಿಳಿಯಲು ಬೇಕು ವೇದಶಾಸ್ತ್ರವನ್ನೋದಲು ಬೇಕು ಭೇದಾಭೇದವ ತಿಳಿಯಲು ಬೇಕು ವೇದಶಾಸ್ತ್ರವ ಓದಲು ಬೇಕು ಭೇದಾಭೇದವ ತಿಳಿಯಲು ಬೇಕು ಸಾಧಿಸಿ ಹರಿಯ ನೆನೆಯಲೇಬೇಕು ಸಾಧಿಸಿ ಹರಿಯ ನೆನೆಯಲೇಬೇಕು ಸಾಧಿಸಿ ಹರಿಯ ನೆನೆಯಲೇಬೇಕು ನರನಾದ ಮೇಲೆ ಹರಿನಾಮ ಹೋ ಹರಿನಾಮ ಹೋ ಹರಿನಾಮ ಜಿಹ್ವೆಯೊಳಿರಬೇಕು ನರನಾದ ಮೇಲೆ ಹರಿನಾಮ ಜಿಹ್ವೆಯೊಳಿರಬೇಕು ನರನಾದ ಮೇಲೆ ಬಂದೆ ರಘುಪತಿ ದಯ ಇರಬೇಕು ಬಂದದ್ದುಂಡು ಸುಖ ಪಡಬೇಕು ಬಂದೆ ರಘುಪತಿ ದಯ ಇರಬೇಕು ದುಂಡು ಸುಖ ಪಡಬೇಕು ತಂದೆ ರಘುಪತಿ ದಯ ಇರಬೇಕು ಬಂದದ್ದುಂಡು ಸುಖ ಪಡಬೇಕು ತಂದೆ ರಘುಪತಿ ದಯ ಇರಬೇಕು ಬಂದದ್ದುಂಡು ಸುಖ ಪಡಬೇಕು ಸಂತತ ಸನ್ಮಾರ್ಗದೊಳಿರಬೇಕು ಸಂತತ ಸನ್ಮಾರ್ಗದೊಳಿರಬೇಕು ಪುರಂದರ ವಿಠಲನ ನೆನೆಯಲೇಬೇಕು ವಿಠಲ. पुरंदर विठ्ठला ಪುರಂದರ ವಿಠಲನ ನೆನೆಯಲೇಬೇಕು ನರನಾದಮೇ. ಹರಿನಾಮ ಜಿಹೆಯೊಳಿರಬೇಕು ನರನಾದ ಮೇಲೆ, ಹರಿನಾಮ ಜಿಹೆಯೊಳಿರಬೇಕು ನರನಾದ ಮೇಲೆ, ಹರಿನಾಮ ಜಿಹೆಯೊಳಿರಬೇಕು ನರನಾದ ಮೇಲೆ, ನರನಾದ ಮೇಲೆ, ನರನಾದ ಮೇಲೆ ಹರಿನಾಮ ಜಿಹೆಯೊಳಿರಬೇಕು ನರನಾದ ಮೇಲೆ, ಹರಿನಾಮ ಹರಿನಾಮ ಹರಿನಾಮ. जय जय अंजनी सुत जय जय देवा हनुमंत, जय जय अंजनी सुत जय जय देवा हनुमंत, जय जय अंजनी सुत जय देवा हनुमंत, जय जय अंजनी सुत जय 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 जय देवा हनुमंत। धन्य धन्य अंजनी सुता, धन्य धन्य अंजनी सुता, धन्य धन्य अंजनी सुता, अंजनी सुता, धन्य धन्य अंजनी सुता, त्याचे नाव हनुमंत, त्याचे नाव हनुमंत, त्याचे नाव हनुमंत। धन्य द्रोणगिरी तो आणिला, द्रोणगिरी तो आणिला, द्रोणगिरी तो आणिला, लक्ष्मणा वाचविला, लक्ष्मणा वाचविला, लक्ष्मणा वाचविला, त्याचे नाव हनुमंत, त्याचे नाव हनुमंत। त्याने सीता शोध केली, त्याने सीता शोध, त्याने भेटविली त्याचे नाव हनुमंत, त्याचे नाव हनुमंत। ऐसा मारुती उपकारी, ऐसा मारुती उपकारी, ऐसा मारुती उपकारी, ऐसा मारुती उपकारी, उपकारी मारुती उपकारी। आ आ आ उपकारी उपकारी, ऐसा मारुती उपकारी, ऐसा मारुती उपकारी। तुका लोळे चरणावरी, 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 त्याचे नाव हनुमंत, त्याचे नाव हनुमंत, त्याचे नाव हनुमंत। धन्य धन्य अंजनी सुता, धन्य धन्य अंजनी सुता, त्याचे नाव हनुमंत, त्याचे नाव हनुमंत, हनुमंत हनुमंत। जय अंजनी सुता, जय जय देवा हनुमंत, जय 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 जय देवा अंजनी हनुमंत, सुता, जय जय देवा हनुमंत, जय जय अंजनी सुता, जय जय देवा, जय जय देवा अंजनी हनुमंत, सुता, जय जय देवा हनुमंत, जय जय हनुमंत, जय जय हनुमंत, जय जय अंजनी सुता, जय जय देवा हनुमंत। जय देव जय देव जय पांडुरंगा, रखुमाई वल्लभ राही वल्लभ भावे जीवलगा। योगी 28 विठवरी उभा, वामांगी रखुमाई दिस दिव्य शोभा। कुंडलिका भेटी पर ब्रह्मालेगा, करणी वाहे भीमा उद्धरी जगा। जय देव जय देव जय देव जय पांडुरंगा, रखुमाई वल्लभ राही वल्लभ पाये शिवलडा। जय देव जय देव। तुळसी माळा गळा कर ठेवून कटी, वासे पीतांबर कस्तुरी ललाटी। देव सुरवर नित्य येती भेटी, गरुड हनुमंत पुढे उभा राहती। जय देव जय देव जय देव जय पांडुरंगा, रखुमाई वल्लभ हे वल्लभ पाये शिवलडा। जय देव जय देव। धन्य वेणुनाद। क्षेत्रपाळा सुवर्णाची कमले पदकमल गळा राई रकुमाबाई राणी सकळा ओवाळू राजा विठोबा सावळा जय देव जय देव जय देव हे पांडुरंगा रकुमाई वल्लभ राईचा वल्लभ आहे शिवराया जय देव जय देव ओवाळू आरत्या कुरवंड्या येती चंद्रभागे माझे सोडून या देती दिंड्या पताका वैष्णव नाचती पंढरीची महिमा वर्णावे कीर्ती जय देव जय देव जय देव जय पांडुरंगा रकुमाई वल्लभ राईचा वल्लभ आहे शिवराया जय देव जय देव आषाढी कार्तिकी भक्त जन येती चंद्रभागे माझे सोडून या देती दिंड्या पताका वैष्णव नाचती पंढरीची महिमा वर्णावे कीर्ती जय देव जय देव जय देव जय पांडुरंगा रकुमाई वल्लभ राहे वल्लभ आहे शिवराया जय देव जय देव योगी 28 विठवरी उभा वामांगी रकुमाई दिस दिव्य शोभा कुंडालिका भेटी परब्रह्मालेका चरणी वाहे भीमा उद्धरी जगा जय देव जय देव जय देव जय पांडुरंगा रकुमाई वल्लभ राईचा वल्लभ पावे जीवनगा जय देव पावे जीवनगा जय देव पावे जीवनगा जय देव जय देव। महदादिदेवा नमो महदादिदेवा नमो महदादिदेव नमो महामहिमने नमो महदादिदेव नमो महामहिमने नमो प्रहलाद वरद ಮೂಲಿಕೆಯ ನರಸಿಂಹ ನರಸಿಂಹ महदादिदेवा नमो महदादिदेवा महदादिदेवा नमो महदादिदेवा नमो। Thank you. ಚಾಚಿ ಚಾಚಿ ಅಡಿಗಡಿಗೆ ಲಂಘಿಸುತ್ತ ಕೋಪದಿಂದ ಸಿಡಿಲಂತೆ ಗರ್ಜಿಸುತ್ತ ನಾಲಗೆ ಚಾಚಿ ಅಡಿಗಡಿಗೆ ಲಂಘಿಸುತ್ತ ಕೋಪದಿಂದ ಮುಗಿ ಬಿಡಿದು ರಕ್ಕಸನ ಕೆಳಗಿನ ಕದಿಂದೊತ್ತಿ ಮುಡಿ ಬಿಡಿದು ರಕ್ಕಸನ ಕೆಳಗಿನ ಕದಿಂದೊತ್ತಿ ಕಡುವುದರ ಬಗೆದೆಯೋ ಕಡುಗಲಿ ನಾರಸಿಂಹ ನಾರಸಿಂಹ ಮಹದಾದಿ ದೇವ ಮಹದಾದಿ ದೇವ ನಮೋ ಮಹದಾದಿ ದೇವ ಮಹದಾದಿ ದೇವ ನಮೋ ಮಹದಾದಿ ದೇವ. ಸರಸಿಯೊಬ್ಬವಹರ ಪುರಂದರಾದಿ ಸಮರ್ಥ ಸುರ ಅಂಬರದಿ ಭೂಮಣಿ ಕರೆಯಲು ಸರಸಿಯೊಬ್ಬವಹರ ಪುರಂದರಾದಿ ಸಮರ್ಥ ಸುರ ಅಂಬರದಿ ಭೂಮಣಿ ಕರೆಯಲು ಸಿರಿ ಸಹಿತ ಗರುಡಾದಿಯಲಿ ನಿಂತು ಭಕ್ತರನು ನಾರಸಿಂಹ ಓಂ ನಮೋ ನಾರಸಿಂಹಾಯ ನಮಃ ನಾರಸಿಂಹ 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 ಸಿರಿ ಸಹಿತ ಗರುಡಾದ್ರಿಯಲಿ ನಿಂತು ಭಕ್ತರನು ಕರುಣಿಸಿದ ಪುರಂದರ ವಿಠಲ ಶ್ರೀ ನಾರಸಿಂಹ ನಾರಸಿಂಹ ಮಹದಾದಿ ದೇವ ಮಹದಾದಿ ದೇವ ನಮೋ ಮಹದಾದಿ ದೇವ ಮಹದಾದಿ ದೇವ ಮಹದಾದಿ ದೇವ ನಮೋ ಮಹದಾದಿ ದೇವ ನಮೋ ಮಹಾಮಣಿಮನೆ ನಮೋ ಪ್ರಹ್ಲಾದ ವರದ ಶ್ರೀಮೂಲಿಕೆಯ ಮಹದಾದಿ ದೇವ ನಮೋ ಮಹದಾದಿ ದೇವ ಮಹದಾದಿ ದೇವ ನಮೋ ಮಹದಾದಿ ದೇವ ಮಹದಾದಿ ದೇವ ಮಹದಾದಿ ದೇವ. गुरुचरणाक वंदन करता गुरुचरणाक वंदन करता गुरुचरणाक वंदन करता हरि मेळेतले गुरु हे अंगेले हरि मेळेतले गुरु हे अंगेले विनयान चरण हे धरता विनयान चरण हे धरता। ನಕ್ಕ ಉಸಿರಾಡು. ಸುತಂಗಿರ ಇಂದ್ರ निर्मल चित्त गोविंद नीने दयालु मंदरोधर अरविंद। ಅರವಿಂದ ಲೋಚನ ನಿನ್ನ ಮಂದರೋಧರ ಅರವಿಂದ ಲೋಚನ ನಿನ್ನ ಮಂದರೋಧರ ಅರವಿಂದ ಲೋಚನ ಲೋಚನ ಆ ಆ ಆ ಆ ಲೋಚನಾರವಿಂದ ಲೋಚನ ಮಂದರೋಧರ ಅರವಿಂದ ಲೋಚನ ನಿನ್ನ ಕಂದೆನೆಣಿಸೋ ಎನ್ನ ನಿನ್ನ ಕಂದನೆಂದೆಣಿಸೋ ಎನ್ನ ನಿನ್ನ ಸಂದೇಹವೇಕಿನ್ನು ಸ್ವಾಮಿ ಮುಕುಂದನೇ ಸಂದೇಹವೇಕಿನ್ನು ಸ್ವಾಮಿ ಮುಕುಂದನೇ ಸಂದೇಹವೇಕಿನ್ನು ಸ್ವಾಮಿ ಮುಕುಂದನೇ ಬಂದೆನ್ನ ಸಲಹೋ ಶ್ರೀ ಬಂದೆನ್ನ ಸಲಹೋ ಶ್ರೀ ಬಂದನ್ನ ಸಲಹೋ ಶ್ರೀ ಪುರಂದರ ವಿಠಲನೆ ನೀನೇ ದಯಾಳು ನಿರ್ಮಲ ಚಿತ್ತ ಗೋವಿಂದ ನೀನೇ ದಯಾಳು ನಿರ್ಮಲ ಚಿತ್ತ ಗೋವಿಂದ ನಿಗಮ ಗೋಚರ ಮುಕುಂದ ಮುಕುಂದ ನಿಗಮ ಗೋಚರ ಮುಕುಂದ ನಿಗಮ ಗೋಚರ ಮುಕುಂದ ನಿಗಮ ಗೋಚರ ಮುಕುಂದ. ಇದೇ ವಿನವು ಮಾಧವ ಮಾಧವ ಸುಧಾಮದಾದಹಿ ಗೋಡವ ಮಾಧವ ಇದೇ ವಿನವು ಮಾಧವ ಮಾಧವ. ಅಂತರ ನಿರ್ಮಲ ಗೋಕುಲ ಶಯನಿಯಾಲೆ ಯಮುನೆ ತೇ ಜಳ ಸ್ವಪ್ನೆ ಸುಂದರ ತರುವರ ದೇವಿ ನವು ಮಾಧವ ಆನಂದಾತ ಸುಂದರ ಗೋಪಿಕಾ ನವು ಮಾಧವ ಮಾಧವ. ಕೃಪೇತಾ ಕರತೋ ಚಾರ ಸ್ವರವೇಣು ನಜರ ಪುರಣತಯಾ ಪುರವ ಮಾಧವ ಇತಿ ವಿನವು ಮಾಧವ ಮಾಧವ ಇತಿ ವಿನವು ಮಾಧವ ವಿನವು ಮಾಧವ ವಿನವು ಮಾಧವ. श्री राम जय राम जय जय राम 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 श्री राम जय राम जय जय। श्री राम जय राम जय जय राम। सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शान्ति शान्ति शान्तिः। ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೆರೆವ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೆರೆವ ದಿವ್ಯ ಗುರುಗಳ ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ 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 ನಮೋ. ವಿದ್ಯಾಧಿರಾಜರ ಕರದಿಂದ ಕುಶಾವತಿ ನದಿ ತೀರದಲ್ಲಿ ಉದಯವಾದ ಜ್ಞಾನದ ಕಡಲು ವಿದ್ಯಾಧೀಶರ ಪಾದ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ. ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಪರಮ ಮಾಡುತ್ತ ಶಮದಮಾದಿಗಳ ಸಾಧನದಿಂದ ರಮಾವಲ್ಲಭನ ಭಕ್ತಿ ಪೂರ್ಣರ ನಮೋ ನಮೋ ಗುರುವರಿಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ವೈರಾಗ್ಯ ನಿಧಿಯ ಪರಮಹಂಸರ ಹರಿಯ ಮಹಿಮೆಯ ತಿಳಿಸಲೆಂದು ಸಕಲ ಸಜ್ಜನರ ಸಲಹಿದೆಂದು ವಿಷ್ಣುದಾಸನು ಶರಣೆಂದು ಮಣಿದನು ಹರಿಗುರು ಚರಣ ಕಮಲಗೆ ನಮೋ ನಮೋ ಗುರುವರಿಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಗುರುವರಿಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ पद्मनाभाले शिष्य इंदिरा तीर्थ महामुनिवर श्री कमलनाथ तीर्थ पद्मनाभाले शिष्य इंदिरा तीर्थ महामुनिवर श्री कमलनाथ तीर्थ कमलनाथाले शिष्य द्वारका तीर्थ द्वारकनाथांगे विद्याधिराजतीर्थ जय जय गोकर्ण मठाधीश। मीराकांताले ग्रंथ भारी सुंदर द्वैत मंडन आणि द्वैतार्थ मंजरी इंदिराकांताले ग्रंथ भारी सुंदर द्वैत मंडन आणि द्वैतार्थ मंजरी संस्कृत साहित्य उत्तम पंडिता संस्कृत साहित्य उत्तम पंडिता शिष्य जनांगेले प्रेम अखंडित शिष्य जनांगेले प्रेम अखंडित जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश। पर्तगाळी कुशामती नैके ते तीरांतु रघुरामचंद्रु श्री विठ्ठलु मठांतु पर्तगाळी कुशामती नैके ते तीरांतु रघुरामचंद्रु श्री विठ्ठलु मठांतु विद्याधिराजाले नित्य पूजनेतु संत श्रीनिवासु सारस्वत उन्नतींतु जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश पर्तगाळी जीवोत्तम तीर्थ द्वारकनाथा तीर्थ विद्याधिराज तीर्थ जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश। विद्याधिराज प्रपत्तिः। विद्याधिनाथं विजयाख्यरामं श्रीविठ्ठलं वीरमनाथनाथं कायेन वाचा मनसा भजन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। वेदान्तसच्छास्त्रपुराणनिष्ठं वेदान्तिनं रामपदाब्जभृङ्गं कारुण्यपूर्णं निजधर्मयुक्तं विद्याधिराजं शरणं विद्याधिराजं शरणं प्रपद्ये। श्रीराघवेन्द्रं परितोषयन्तं श्रीशप्रियं सद्गुणशीलवन्तं तं पर्तगाळी सुयतिं गुणाढ्यं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। भूक्रोडभक्तं गुरुपुङ्गवन्तं स्मेराननं निर्मलशुद्धगात्रं विद्यार्थिसंसेयपदारविन्दं तं योगिवर्यं पापेभ्यः च प्रतिग्रहात् सद्यः प्रहति सर्वदुष्कृतं तत्पावमानि वीरहं पोनामि। क्रय विक्रयात् योनिदोषात् भक्त्यात् भोज्यात् प्रतिग्रहात् असंभोजनाच्चापि नृशंसं तत्पावमानिभिरहं पुनामि। दुर्याष्टं दुराधीतं पापं यच्चाजानतो कृतं। अयाजिताश्च संयाज्यास्तत्पावमानिभिरहं पुनामि। अमन्त्रमन्नं यत्किञ्चिद्धूयते च हुताशने संवत्सरकृतं पापं तत्पावमानिभिरहं पुनामि। मृतस्य यो न यो मृतस्य धाम विश्वा देवेभ्यः पुण्यगन्धाः तान् आपः प्रवहन्तु पापं शुद्धा गच्छामि सुकृतामुलोकम्। तत्पावमानिभिरहं पुनामि। ॐ पावमानि स्वस्त्ययरीर्गाभिर्गच्छति नान्दनं पुण्यां च भक्ष्यान् भक्षयत्यमृतत्वं च गच्छति। पावमानि पितॄन् देवान् ध्यायेद्यश्च सरस्वतीं पितॄं तस्योपवर्ते तत्क्षीरं सर्पिर्मधोदकम्। पावमानं परं ब्रह्म शुक्रं ज्योतिः सनातनं ऋषिं तस्योपतिष्ठे तत्क्षीरं सर्पिर्मधोदकम्। पावमानं परं ब्रह्म ये पठन्ति मनीषिणः सप्तजन्म भवेद् विप्रो धनाढ्यो वेदपारगः। दशोत्तराण्यऋचांश्चैव पावमानि शतानि शत। एतज्जुहञ्जपेन्मन्त्रं घोरमृत्युभयं हरेत्। एतत्पुण्यं पापहरं रोगमृत्युभयापहं पठतां शृण्वतां चैव ददाति परमां गतिं। शतधारमुत्समक्षीयमाणं विपश्चितं पितरं वक्त्वानां मेलिं मदन्तं पित्रोरुपस्थेतुं रोचति बिभृतं सत्यवाचम्। ऋचो अक्षरे परमे व्योमन्यस्मिन् देवा निषेदुः यस्तन्न वेद किमृचा करिष्यति इत्तद्विदुस्त इमे समासते। ओमतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः। इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य वांसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः। अतो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पश्यते। इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः। दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जाग्रवांसस्समिन्धते विष्णोर्यत् परमं पदम्। दोघ लोक बसा। ओम दोघ लोक बसले। ओम ओम नमो नारायणाय स्वाहा। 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 नारायणाय इदं नमः एकलो। ओम ब्रह्मणे नमः स्वाहा। ओम विनायकाय नमः स्वाहा। ओम दुर्गायै नमः स्वाहा। ओम क्षेत्रपालाय नमः स्वाहा। ओम वायवे नमः स्वाहा। ओम अंतरिक्षाय नमः स्वाहा। ओम अश्विभ्यां नमः स्वाहा। ओम इंद्राय नमः स्वाहा। ओम अग्नये नमः स्वाहा। ओम यमाय नमः स्वाहा। ओम निर्ऋतये नमः स्वाहा। ओम वरुणाय नमः स्वाहा। ओम वायवे नमः स्वाहा। ओम सोमाय नमः स्वाहा। ॐ ईशानाय नमः स्वाहा। ॐ ब्रह्मणे नमः स्वाहा। ॐ सोमाय नमः स्वाहा। ॐ ईशानाय नमः स्वाहा। ॐ इन्द्राय नमः स्वाहा। ॐ अग्नये नमः स्वाहा। ॐ यमाय नमः स्वाहा। ॐ निर्ऋतये नमः स्वाहा। ॐ वरुणाय नमः स्वाहा। ॐ वायवे नमः स्वाहा। ॐ अष्टवसुभ्यो नमः स्वाहा। ॐ एकादशरुद्रेभ्यो नमः स्वाहा। ॐ द्वादशादित्येभ्यो नमः स्वाहा। ॐ अश्विभ्यां नमः स्वाहा। ॐ विश्वेभ्यो देवेभ्यः स्वाहा। ॐ सप्तयक्षेभ्यो नमः स्वाहा। ॐ भूतनागेभ्यो नमः स्वाहा। ॐ गन्धर्वाप्सरोभ्यो नमः स्वाहा। ॐ स्कन्दाय नमः स्वाहा। ॐ नन्दीश्वराय नमः स्वाहा। ॐ शूलाय नमः स्वाहा। ॐ महाकालाय नमः स्वाहा। ॐ दक्षाय नमः स्वाहा। ॐ दुर्गायै नमः स्वाहा। ॐ विष्णवे नमः स्वाहा। ॐ स्वधायै नमः स्वाहा। ॐ मृत्युरोगेभ्यो नमः स्वाहा। ॐ गणपतये नमः स्वाहा। ॐ अद्भ्यो नमः स्वाहा। ॐ मरुद्भ्यो नमः स्वाहा। ॐ पृथिव्यै नमः स्वाहा। ॐ गङ्गादिनदीभ्यो नमः स्वाहा। ॐ सप्तसागरेभ्यो नमः स्वाहा। कोन्ने उल्लोचना उल्लोचना। ॐ मेरवे नमः स्वाहा। ॐ गदायै नमः स्वाहा। ॐ त्रिशूलाय नमः स्वाहा। ॐ वज्राय नमः स्वाहा। ॐ शक्तये नमः स्वाहा। ॐ दण्डाय नमः स्वाहा। ॐ खड्गाय नमः स्वाहा। ॐ पाशाय नमः स्वाहा। ॐ अङ्कुशाय नमः स्वाहा। ॐ गौतमाय नमः स्वाहा। ॐ भरद्वाजाय नमः स्वाहा। ॐ विश्वामित्राय नमः स्वाहा। ॐ कश्यपाय नमः स्वाहा। ॐ जमदग्नये नमः स्वाहा। ॐ वसिष्ठाय नमः स्वाहा। ॐ अत्रये नमः स्वाहा। ॐ अरुन्धत्यै नमः स्वाहा। ॐ ऐन्द्रियै नमः स्वाहा। ॐ कौमार्यै नमः स्वाहा। ॐ ब्राह्म्यै नमः स्वाहा। ॐ वाराह्यै नमः स्वाहा। ॐ चामुण्डायै नमः स्वाहा। ॐ वैष्णव्यै नमः स्वाहा। ॐ माहेश्वर्यै नमः स्वाहा। ॐ वैनायक्यै नमः स्वाहा। ॐ ॐ नमो नारायणाय स्वाहा। ॐ पंपरदेवतायै नमः स्वाहा। ॐ गुरुभ्यो नमः स्वाहा। ॐ संसर्वदेवताभ्यो नमः स्वाहा। ॐ संसर्वगुरुभ्यो नमः स्वाहा। ॐ गङ्गरुडाय नमः स्वाहा। ॐ वें वेदव्यासाय नमः स्वाहा। ॐ दुन्दुर्गायै नमः स्वाहा। ॐ संसरस्वत्यै नमः स्वाहा। ॐ धर्माधिपतयो यं यमाय नमः स्वाहा। ज्ञानाधिपतये वां वायवे नमः स्वाहा। वैराग्याधिपतये शिं शिवाय नमः स्वाहा। ऐश्वर्याधिपतये इं इन्द्राय नमः स्वाहा। अधर्माधिपतये निन्निरतये नमः स्वाहा। ॐ अज्ञानाधिपतये दुन्दुर्गायै नमः स्वाहा। ॐ अवैराग्याधिपतये काङ्कामाय नमः स्वाहा। ॐ अनैश्वर्याधिपतये रुं रुद्राय नमः स्वाहा। ॐ पंपरमपुरुषाय नमः स्वाहा। ॐ आधाररूपिण्यै शं शक्त्यै नमः स्वाहा। ॐ वां वायुकूर्माय नमः स्वाहा। ॐ अम्मनन्ताय नमः स्वाहा। ॐ ब्रह्मपृथिव्यै नमः स्वाहा। ॐ क्षीं क्षीरसागराय नमः स्वाहा। ॐ श्वें श्वेतद्वीपाय नमः स्वाहा। ॐ दिं दिव्यरत्नात्मकमहामण्डपाय नमः स्वाहा। ॐ पं पद्माय नमः स्वाहा। ॐ सूर्यमण्डले नारायणाय नमः स्वाहा। सोममण्डले विष्णवे नमः स्वाहा। हुताशनमण्डले नान्नारसिंहाय नमः स्वाहा। सत्त्वाभिमानिन्यै श्रीं श्रियै नमः स्वाहा। रजोभिमानिन्यै दुन्भूं भूम्यै नमः स्वाहा। तमोभिमानिन्यै दुन्दुर्गायै नमः स्वाहा। ॐ आमात्मने नमः स्वाहा। ॐ अन्तरात्मने नमः स्वाहा। ॐ पं परमात्मने नमः स्वाहा। ॐ ज्ञां ज्ञानात्मने नमः स्वाहा। ॐ विं विमलायै नमः स्वाहा। ॐ उं उत्कर्षिण्यै नमः स्वाहा। ॐ ज्ञां ज्ञानायै नमः स्वाहा। ॐ क्रीं क्रियायै नमः स्वाहा। ॐ यों योगायै नमः स्वाहा। ॐ ब्रं ब्रव्यै नमः स्वाहा। ॐ संसत्यायै नमः स्वाहा। ॐ ईमीशानायै नमः स्वाहा। ॐ अम् अनुग्रहायै नमः स्वाहा। योगपीठस्वरूपात्मने अम् अनन्ताय नमः स्वाहा। ॐ ॐ नमो नारायणाय स्वाहा। ॐ लं लक्ष्म्यै नमः स्वाहा। ॐ धन्धरायै नमः स्वाहा। ॐ कृङ्कृद्धोलकाय नमः स्वाहा। ॐ तं सहस्रोलकाय नमः स्वाहा। ॐ मं महोलकाय नमः स्वाहा। ॐ तं सहस्रोलकाय नमः स्वाहा। ॐ वीं विरोलकाय नमः स्वाहा। ॐ तं सहस्रोलकाय नमः स्वाहा। ॐ जुञ्जुलकाय नमः स्वाहा। ॐ तं सहस्रोलकाय नमः स्वाहा। ॐ वां वासुदेवाय नमः स्वाहा। ॐ मां मायायै नमः स्वाहा। ॐ सं सङ्कर्षणाय नमः स्वाहा। ॐ जञ्जयायै नमः स्वाहा। ॐ प्रम्प्रद्युम्नाय नमः स्वाहा। ॐ कृङ्कृत्यै नमः स्वाहा। ॐ अम्मनिरुद्धाय नमः स्वाहा। ॐ शां शान्त्यै नमः स्वाहा। ॐ क्लीं केशवाय नमः स्वाहा। Thank you. कामानां समर्दयित्रे सर्वानः कामान् समर्दय स्वाहा। इष्टकृते अग्नय इदं मम त्रिसन्धानऋद्विग्रन्थिं विसृज्य ॐ रुद्राय पशुपतये स्वाहा। पशुपते रुद्राय इदं मम अपौपसृज्य अयाश्चयान्ति प्रायश्चित्ताद्योः ॐ अयाश्चाग्निश्च नधिशस्ति च सत्यमि त्वमया असि अयसा वयसा कृतो यासं हव्यमुषे यानो देवेश अयासे अग्नय इदं मम अतो देवा कामो मेधातिथिर्देवा गायत्री प्रायश्चित्ताद्योः ॐ अतो देवा भवन्तु नो यतो विष्णुर्यक्रमे पृथिव्या सप्तधामभिः स्वाहा। देवेभ्यः इदं नमः इदं विष्णुः कामो मेधातिथिर्देवा गायत्री प्रायश्चित्ताभिराज्योः ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पांसुरे स्वाहा। विष्णव इदं मम यस्य समस्तव्याप्तीनां विश्वामित्र भृगुभृत्पाज प्रजापृषय अग्निवायु सूर्य प्रजापतियो देवता गायत्रिष्णुर्दुन्नाम्भि प्रायश्चित्ताद्यहोमे नियोगः ॐ भूः स्वाहा अग्नये अनिरुद्धाय इदं मम ॐ भुवः स्वाहा वायवे प्रद्युम्नाय इदं मम ॐ स्वस्वाहा सूर्याग्ने सङ्कर्षणाय इदं मम ॐ भूर्भुवः स्वस्वाहा प्रजापते श्री वासुदेवाय इदं मम ततो ब्रह्म सप्ताद्याहुतिं घोष्यामि ॐ अयाचाग्निश्च नभिशस्ति च सत्यमि त्वमया असि अयासा वयसा कृतो यासं हव्यमुह्ये यानो देवेषजं स्वाहा। अयासे अग्नये नमः ॐ अतो देवा भवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा। देवेभ्यः इदं नमः ॐ इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पांसुरे स्वाहा। विष्णवै नमः ॐ भूः स्वाहा ॐ भुवः स्वाहा वायवे प्रद्युम्नाय नमः ॐ स्वस्वाहा सूर्याग्ने सङ्कर्षणाय नमः ॐ भूर्भुवः स्वस्वाहा प्रजापते श्री वासुदेवाय नमः। अनाज्ञातमिति मन्त्रद्वयस्य हिरण्यगर्भोऽग्निरनुष्टुप ज्ञाता ज्ञातदोषनिबर्हणार्थं प्रायश्चित्ताद्यहोमे नियोगः ॐ अनाज्ञातं यदा ज्ञातं यज्ञस्य क्रियते मिथो अग्ने तदस्य कल्पयत्विधिवेत्थ यथा तथा स्वाहा। अग्नय इदं मम ॐ पुरुषः संमितो यज्ञो यज्ञः पुरुषसंमितः अग्ने तदस्य कल्पयत्वधिवेत्थ यथा तथा स्वाहा। अग्नय इदं मम ॐ यत्पाकत्रेत्याप्यस्तृतो मे प्रायश्चित्ताद्यहोमे नियोगः ॐ यत्पाकत्रामनसा यद्धीनदक्षाणयज्ञस्य मन्वते मत्यासः अग्निष्टद्धोता ऋतुविद्वीरामयदिष्ठो देवामृतिनो यजाति स्वाहा। अग्नय इदं मम ॐ यदो देवा अभितपामृतसृटुप मन्त्र तन्त्र विपर्यासाय प्रायश्चित्ताद्यहोमे नियोगः ॐ यद्वो प्रयूति देवहेळनम् रायो अस्माभिदुच्चुनायते यत्रात्मन्मरुतस्तन्निधेतन स्वाहा। मरुद्भ्य इदं मम आचार्यः साङ्गता सिद्ध्यर्थं सर्वप्रायश्चित्तं करिष्ये ॐ भूर्भुवः स्वः स्वाहा। प्रजापत्यात्मने श्रीवासुदेवाय इदं मम आपो ज्योतिरसोमृतं ब्रह्म भूर्भुवस्वरों पूर्वोक्त एवं गुणविशेषेण विशिष्टायां शुभपुण्यतिथौ श्रीमन्मध्वाचार्याणां हृत्कमलमध्ये निवासी अनन्तकल्याण गुणपरिपूर्णक्षीराब्धिशायी श्रीविष्णुप्रेरण्या शृणुप्रीत्यर्थं मया आचार्यादि ब्राह्मणद्वारा आचरित लघुविष्णु जपहोम विधानस्य संपूर्ण फल प्राप्त्यर्थं सर्वकर्म प्रपूरणीं भद्र द्रव्यदां पूर्णाहुतिम् आज्येन होष्यामि। अग्न्यन्तर्थे यत्र अधवरा ॐ यज्ञन्तर्गत पर ॐ अग्ने त्वं मृडनामासि मृडाग्नये नमः ध्यायामि मृडाग्नये नमः गन्धं समर्पयामि मृडाग्नये नमः माल्यार्थे पुष्पं समर्पयामि मृडाग्नये नमः स्वाहा स्वधाभ्यां नमः हरिद्रां कुङ्कुमं समर्पयामि। मृडाग्नये नमः। धूपदीपार्थे अक्षतान्तमर्पयामि। नैवेद्यार्थे स्थापितघृतोपहारनैवेद्यम्। ॐ प्राणात्मने नारायणाय स्वाहा। ॐ अपानात्मने वासुदेवाय स्वाहा। ॐ व्यानात्मने सङ्कर्षणाय स्वाहा। ॐ उदानात्मने प्रद्युम्नाय स्वाहा। ॐ समानात्मने श्री अनिरुद्धाय स्वाहा। नैवेद्यं समर्पयामि। नैवेद्यमध्ये पानीयम् उत्तरापोषणं हस्तप्रक्षारणं मुखप्रक्षारणं करोद्वर्तनार्थे चन्दनं मुखवासार्थे पूगीफलताम्बूलदक्षिणां नीराजनं समर्पयामि। ॐ अग्निन्दूतं वृणीमहे होतारं विश्ववेरसम् अस्य यज्ञस्य सुकृतं मन्त्रपुष्पाञ्जलिं समर्पयामि। अनेन मृडाग्निपूजनेन भगवान् यज्ञन्तर्गतपरशुरामः प्रीयतां प्रीतो भवतु। तत्सत् श्रीकृष्णार्पणमस्तु। तुम्ही आजी संकल्प केलं तसले हे लघुविष्णू विधानांची पूर्णाहुती आता जाता। सर्व हविस्सु तुम्ही अर्पण केल्लो आत्ता संपूर्णतेचो हो संदर्भ देवा लागीं प्रार्थना करूंक या। फलम अभिघार्य ओम श्री केशवाय नमः। ओम नारायणाय नमः। ओम माधवाय नमः। ओम गोविंदाय नमः। ओम विष्णवे नमः। ओम मधुसूदनाय नमः। ओम त्रिविक्रमाय नमः। ओम वामनाय नमः। ओम श्रीधराय नमः। ओम ऋषिकेशाय नमः। ओम पद्मनाभाय नमः। ओम दामोदराय नमः। ओम सम पाय जोड सुनराबा दोन्ही पाय जोड सुनराब का यजमानान। ओम इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सफलावाप्तिर्भवेत् जन्मनि जन्मनि। दोन्ही हातान घाल का। ओम फलेन फलितं सर्वं त्रैलोक्यं सचराचर तस्मात् फलप्रदानेन सफलाश्च मनोरथाः। ओम याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वं हसः। ओम युवं वस्त्राणि पिबसावसाथे युवोरछिद्रामन्तोहसर्गाः अवातिरतमन्द्रतानि विश्वरतेन मित्रावरुणा सचेथे। यज्ञनारायणाय नमः। फलं समर्पयामि। समुद्रादुर्मृत्येकादर्श सूक्तस्य वामदेव आपो जगति पूर्णाहुति होमे विनियोगः। हरिः ॐ समुद्रादूर्मिर्मधुमामुदारदुपांशुना सममृतत्वमानट घृतस्य नाम गुह्यं यजते जिह्वा देवानाममृतस्य नाभिः वयं नाम प्रब्रवाम घृतस्यात्मेन यज्ञे धारयामा नमोभिः उपब्रह्मा शृण्वच्छस्य मानं चतुशृङ्गोऽवमीद् गौर एतत् चत्वारि शृङ्गात्रयोऽस्य पादा द्वे शीर्षे सप्तस्तासोऽस्य त्रिधा बद्धो वृषभोरोरवीति महो देवो मर्त्याम् आविवेश त्रिधा हितं पणिभिर्गुह्यमानं गवी देवासो घृतमन्वविन्दन् इन्द्र एकं सूर्य एकं जजानवेनादेकं स्वधया निष्ठतक्रतोः एता अर्हन्ति हृद्यात् समुद्राच्छतव्रजारि पुनानावचक्वे घृतस्य धाराभिजाकशीमि हिरण्ययो वेतसो मध्यासां सम्यक् स्रवन्ति सरितो नधेना अन्तर्हृदा मनसा पूयमानाः एते अर्हन्त्यूर्मयो घृतस्य मृगा इव क्षिपणोरिकमानाः सिन्धोरिव प्राध्वनेषु घनासो व्यातः प्रमय पतयन्ति यौहाः घृतस्य धारा अरुषो न वाजी काष्ठा भिन्दन्नूर्मिभिः पिन्वमानः अभिप्रवन्त समानेव योषाः कल्याण्यास्मयो मानासो अग्निं घृतस्य धारा समिधो न सन्तताजुषाणो हरीयति जातवेदाः कन्या इव वहतु मे तवावु अन्यं जाना अभिचाकशीमि यत्र सोमः सूयते यत्र यज्ञो घृतस्य धाराम् अभितत्पवन्ते अभ्यर्हत सुष्ठुतिं गव्यमाजीमस्मासु भद्रा द्रवीणानि दत्ता। इमै यज्ञन्नायत देवतानो घृतस्य धारा मधुमत्पवन्ते धामन्ते विश्वं भुवनमधिश्रितमन्तः सामुद्रे हृद्यान्तरायुषे अपामनीके समिथे याभृतस्तमश्याम मधुमन्दन्त ऊर्मिं स्वाहा। म्हणा अद्भ्य इदन्न मम ओम विद्योतिषा बृहता भात्यग्निराविर्विश्वानि कृणुते महित्वा प्रादेवीर्माया सह ते दुरेवाशिषीते शृङ्गे रक्षसे विनिक्वे स्वाहा। अग्नय ओम विश्वेभ्यो देवेभ्यः स्वाहा। म्हणा विश्वेभ्यो देवेभ्यः इदं न मम। तशी उजवी दिकाने प्रदक्षिण काढून नमस्कार करा। ओम अग्नेन सुपथा राये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यास्मज्जुहुराणमेनो भूयिष्ठां ते नम उक्तिं विधेमा। यजमान एकदा मुशे बर्हिषि पूर्णपात्रं निनयेत चौकस। पूर्णमसि पूर्णं मे भूयाः सुपूर्णमसि सुपूर्णं मे भूयाः सदसि सन मे भूयाः सर्वमसि सर्वं मे भूयाः अक्षत्रसि मां मे क्षेष्ठाः प्राच्यां दिशि देवारत्विजो मार्जयन्तां दक्षिणस्यांसि मासा पितरो मार्जयन्ताम् अप उपस्पृश्य प्रतीच्यां दिशि ग्रहाः पशवो मार्जयन्ताम् उदीच्यां दिश्यापोषधे वनस्पतयोर्मार्जयताम् ऊर्ध्वायां दिशि यज्ञः संवत्सरः प्रजापतिर्मार्जयन्ताम् आपो अस्मानित्यस्य देवश्रवा आपस्तु मार्जने विनियोगः। ओम आपो अस्मान् मातरः शुन्धेन्तु घृतेन नोग्धपवः पुनन्तु विश्वं हिरिप्रं प्रवहन्ति देवी रुजिराभ्यः शुचिरा पूतये मे। इदमापः सिन्धुद्वीप आपोऽनुष्टुपमार्जने विनियोगः। ओम इदमापः प्रवहत यत्किञ्च दुरितं मयि यद्वाहमभिदुद्रोह यद्वाशेप उतानृतं सुमित्र्यान आपोषधयः सन्तो दुर्मित्र्यास्तस्मै सन्तो योऽस्मान् वेष्टि यञ्च वयं दिश्मः तं हन्मे निरतिदेशे कुशाग्रैरपस्यञ्चेत। ओम माहं प्रजां परासिचयानस्या वरिस्तना समुद्रे वो निनयानि स्वम्पाथो अपीथ। मणा भागीरथी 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 गंगा गंगेति यो ब्रूयात् यो जनानां शतैरपि मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। परिस्तरणानि उत्तरे विसृजेत। अग्नेः परिसमूहनं पर्युक्षणम्। यजमानान पहिले वारी बशे। ओम विश्वानिनो दुर्गः जातवेदः सिन्धुन्ननावादुरिताति पर्हि। ओम अग्नेय त्रिवन्नमसा गृणानः। ओम अस्माकं बोध्यविता तनूनाम्। ओम यस्मारदाकीर्णामन्यमानः। ओम अमर्त्यं मर्त्योजो हविमे जातवेदो यशोऽस्मासु धेहि प्रजाभिरग्निमृतत्वमवश्यां यस्मै त्वं सुकृते जातवेदौ लोकमग्ने कृणवस्योनम् अश्विनं सपुत्रिणं वीरवन्तं गोमन्तं रयिन्नाशते स्वस्ति। अग्नये नमः। गन्धं समर्पयामि, पत्रं समर्पयामि, पुष्पं समर्पयामि, धूपदीपार्थे अक्षतान् समर्पयामि, नैवेद्यार्थे स्थापित नैवेद्यम्। ओम प्राणाय स्वाहा, ओम अपानाय स्वाहा, ओम यानाय स्वाहा, ओम उदानाय स्वाहा, ओम समानाय स्वाहा। नैवेद्यं समर्पयामि। नैवेद्यमध्ये पानीयम् उत्तरापोषणमस्तप्रक्षारणं मुखप्रक्षारणं करोद्वर्तनार्थे चन्दनं मुखवासार्थे पूगीफलताम्बूलदक्षिणां नीराजनं समर्पयामि। ओम अग्निस्तु विश्रवत्तमं तु विब्रह्माणमुत्तमम् अतूर्त्वं श्रावयत्पतिं पुत्रं ददाति दाशुषे। अग्नये महामन्त्रपुष्पाञ्जलिं समर्पयामि। अग्ने त्वन्न इति गौपायनालौपायना बन्धुः सुबन्धुर्विप्रबन्धुश्चैकरचारकः अग्निर्देवता द्विपदा विराट् छन्दः अग्न्युपस्थाने विनियोगः। ओम अग्नये त्वन्नो अन्तमवतत्राता शिवो भवावरोध्याः वसोरग्निर्वसुश्रवाच्छानक्षिद्विमत्तमं रयिन्दाः सनो बोधिश्रुधियवमृक्षाणो अगायतत्समस्मात् तन्त्वा शोचिष्टदीदिव सुम्नाय नूनमीमहे सखिभ्यः। परशुरामाय नमः। प्रार्थनां समर्पयामि। ओं च मे स्वरश्च मे यज्ञोपजते नमश्च यत्ते नूनं तस्मै त उपयत्ते अतिरिक्तं तस्मै ते नमः। अग्नये नमः। यजमानीन यजमान हात लावचो यजमानान म्हणचे ओम स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं। तेज आरोग्यं देहि मे हव्यवाहन देहि मे हव्यवाहन देहि मे हव्यवाहनाय नमो नमः। भटमामान सांगेल तशी करा, तुम्ही गोत्राने सांगा। आत्रियार्चनानुसजावाश्वरी त्रिप्रभराम त्रिगोत्रोत्पन्न मुकुंद शर्मा अहं भो अग्ने त्वां म्हणा, भो अग्ने त्वाम् अभिवादयामि, भो अग्ने त्वाम् अभिवादयामि, भो अग्ने त्वाम् अभिवादयामि। कुत्सो मानस्तु केति कुत्सो रुद्रो जगति विभूतिग्रहणे विनियोगः। ॐ मानस्तोकेतन ये मान आयौ मानो घोषु मानो अश्वेशुरीरुषः वीरान् मानो रुद्रभामितो वधीर् हविष्मन्तः सदमित्वा हवामहे। कश्यपस्य त्र्यायुषमिति कण्ठे अगस्त्यस्य त्र्यायुषमिति नाभौ यद्देवानां त्र्यायुषमिति दक्षिणस्कन्धे उज्वखन्दे तन्मे अस्तु त्र्यायुषमिति वामस्कन्धे सर्वमस्तु शतायुषमिति शिरसि धारयेत। पवित्र कडा तेज बटाक विभूत लांब घेया, तुमगेले यजमान इले मागेले या। हात धुवून घेया, पवित्र घालून घेया। यस्य स्मृत्या च नामोक्त्या तपोयज्ञक्रियारिषु न्यूनं संपूर्णता याति सद्ये वन्दे सद्यो वन्दे च मच्युतं मन्त्रन्यूनं क्रियाहीनं भक्तिहीनं जनार्दन यत्कृतं तु मया देव परिपूर्णं तदस्तु मे। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयेत त अनेन। मया म्हणा संकल्पित मम जन्मनः सकाशात् अथवा मम पूर्वजानां कृत कायिक वाचिक मानसिक ज्ञात अज्ञात रहसि प्रकाशे कृतानां पापानां निमित्तेन अस्मिन् संसारे संभावित नानाविध आपत्ति विपत्ति रोगबाधा विघ्न कष्ट दुःख चिंता दुस्वप्न दुष्शकुन अपमृत्यु आदि नानाविध क्लेशानां निरसन अर्थं सकल पाप परिहारकर्ता पुण्यप्रदाता मुख्यप्राण अंतर्गत श्री महाविष्णोः प्रसाद सिद्धि पूर्वकं मनसि चिंतित सकल कार्येषु उत्तरोत्तर यश विजय सुख संपत् भवनादि इष्ट सिद्ध्यर्थं कष्ट परिहारार्थं समस्त सन्मंगल प्राप्ति कामः अद्य आचरित लघुविष्णु महायज्ञेन भगवान यज्ञ अंतर्गत श्री परशुरामः प्रीयतां प्रीतो भवतु। तत्सत् श्री कृष्णार्पणमस्तु। तुम्ही सकाळ धोरणो देवालयात राग बसून केलेलं तसलं यज्ञ अनेक देवपूजा कसं तुम्ही केली नस पळे ते पुरा यत्करोषि यदश्नासि यज्ञहोसि ददासि यत् यत्तपस्यसि कौंतेय तत्कुरुष्व मदर्पणं कृष्णार्पण म्हळ्यार परमात्माला सन्निधींतू सीधा वचून पावत खंय ते तत्फल तुमकां तो देव महाविष्णू अनुग्रह करता। आचार्यः आवाहितदेवतानां प्रसन्नपूजनं च करिष्ये। अथ ध्यानम् उद्यद्भास्वत्समाभासश्चिदानन्देकदेहवान् चक्रशङ्खगदापद्मधरोऽध्येयोऽहमीश्वरः लक्ष्मीधराभ्यां मात्लिष्टसुमूर्तिगणमध्यकः ब्रह्मवायुशिवायीश विपैश्चक्रादिकैरपि सेव्यमानोऽधिकं भक्त्या नित्यनिःशेषिशक्तिमान् मूर्तयुष्टाविध्येयाश्चक्रशङ्खवराभयैः युक्ताः प्रदीपवर्णाश्च सर्वाभरणभूषिताः। श्रीमहाविष्णवे नमः। ध्यायामि। ॐ श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ प्रीत्यर्थं प्रतिगृह्यतां गन्धं समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यतां पुष्पं समर्पयामि। धूपदीपार्थे अक्षतान् समर्पयामि। नैवेद्यार्थे स्थापित पञ्चखर्जूरादिनैवेद्यं निवेदयामि। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यन्त्वर्तेन परिहिञ्चामि। ॐ नमो नारायणाय। ॐ वन्दे वन्द्यं सदानन्दं वासुदेवं निरञ्जनम् इन्दिरापतिमाद्यादिवरदेशवरप्रदं नमामि निखिलाधीश किरीटागृष्टपीठवत् हृत्तमशमनेर्काभं श्रीपतेः पादपङ्कजं जाम्बूनदाम्बराधारं नितम्बं चिन्त्यमेहितुः स्वर्णमञ्जीरसंवीतम् आरूढं जगदम्बया। श्रीमहाविष्णवे नमः। स्थापितनैवेद्यं समर्पयामि। नैवेद्यमध्ये पानीयम् उत्तरापोषणं हस्तप्रक्षालनं मुखप्रक्षालनं करोद्वर्तनार्थे चन्दनं मुखवासार्थे पूगीफलताम्बूलं पूजा षाड्गुण्यार्थं हिरण्यपुष्पदक्षिणां समर्पयामि। श्री ये जाति यजमान उठान रबा हां देवा पांय पण रबा आरती जाता। ॐ श्रिये जात श्रिया निरीयाय श्रियं वयो जरितृभ्यो ददाति श्रियं वसानामृतत्वमायन् भवन्ति सत्या समिथामि तद्रौ श्रिय एव एनन्तच्छ्रियामा ददाति सन्ततमृचावषट्कृत्यं सन्तत्यै सन्धीयते प्रजया पशुभिर्य एवं वेद। ॐ कोटयो ब्रह्महत्यानामगम्यागम्य कोटयः दहत्यालोकमात्रेण विष्णोस्सारार्तिकं मुखम्। ॐ नमो महद्भ्यो नमो अर्भकेभ्यो नमयवभ्यो नमाचनेभ्यः यजाम देवान्यदेशक्रमामुमाज्याय शक्ष्यं तुमावृक्ष्य देवाः। ॐ ममत्तु नः परिजमावतरः ममत्तु वातो अपामृहण्णमान् शिशीतमिन्द्रापर्वतायुवन्नस्तन्नो विश्वे वरिवस्यन्तु देवाः। कथा ते अग्ने शुचयन्त आयोर्दधाचुर्वाजेभिराजुचाणाः उभे यत्तोकेतन येरधानामृतस्य धाम निर्णयन्त देवाः। ॐ यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। यजमान पवित्र कडा पवित्र काण आरती घ्या। आरती घेतल्यानंतर हात धुवून परत पवित्र घालून घ्यायचे। ॐ राजाधिराजाय प्रसह्य साहिने नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायी स्यात् सार्वभौमः सार्वायुषान्तादापरार्धात् पृथिव्यै समुद्रपर्यन्ताया एकराळिति तदप्येष श्लोकोऽभिहितो मरुतः परिवेष्टारो मरुत्तस्यावसन् गृहे आविक्ष्य तस्य कामप्रेर्विश्वे देवाः सभासद इति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। म्हणा विद्या बुद्धी धनैश्वर्य पुत्र पौत्रादि संपदः पुष्पांजलि प्रदानेन देहि मे ईप्सितं वरं। महाविष्णवे महामंत्रपुष्पांजलिं समर्पयामि। तवळच्या वरी प्रदक्षिण काढून नमस्कार करा। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणं पदे पदे। पापोऽहं पापकर्माहं पापात्मा पापसंभवः त्राहि मां कृपया देव शरणागतवत्सल। प्रदक्षिण नमस्कारान् समर्पयामि। छत्रादि सर्वे राजोपचारार्थे अक्षतान् समर्पयामि। हस्ते पुष्पाक्षतान् गृहीत्वा प्रार्थयेत। म्हणा गतं पापं गतं दुःखं उट्टू लोकांना म्हणून चेडना गतं दारिद्र्यं एव च आगताः सुख संपत्तिः पुण्योऽहं तव दर्शनात् ऋण रोगादि दारिद्र्य पापक्षुत अपमृत्यवः भय शोक मनस्तापा नश्यन्तु मम सर्वदा न क्रोधः न च मात्सर्यं न लोभः नाशुभामतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे कर्मणा मनसा वाचा याचेष्टा मम नित्यशः केशवाराधने सा स्यात् जन्म जन्मान्तरेष्वपि। श्री महाविष्णवे नमः। प्रार्थनां समर्पयामि। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयेत अनेन आवाहितदेवतानां पञ्चोपचारप्रसन्नपूजनेन भगवान् मुख्यप्राणान्तर्गत श्री महाविष्णुः प्रीयतां प्रीतो भवतु। तत्सच्छ्रीकृष्णार्पणमस्तु। ब्राह्मणद्वारा कृतजपहोम श्रेयो ग्रहणं करिष्ये। श्रेयः शान्तिरस्तु पुष्टिरस्तु शान्तिः पुष्टिस्तुष्टिश्चास्तु। भवन्नियोगेन त्वया सङ्कल्पित श्री सीतापति रामचन्द्र वीरविठ्ठलसन्निधौ सङ्कल्पित लघुविष्णुविधानाङ्गत्वेन अन्यब्राह्मणसहाय्येन कृत जप होमस्य पूजाविधानासि यज्ञकर्मणि अन्यब्राह्मणसहाय्येन कृत आचार्यत्वेन च यज्जन्यं श्रेयः तत्तुभ्यं दास्ये। तेन त्वम् आयुष्मान् आरोग्यवान् पुण्यवान् कल्पोक्तफलवान् भव। सकाळी तुम्ही दिलील तसल हे तुम्ही भटमामाला विनंती केली। अस्य यागस्य निष्पत्तौ भवन्तः अभ्यर्थिता मया सुप्रसन्नैश्च कर्तव्यं कर्मेदं विधिपूर्वकं सुम्मे विनंती केली भटमामाले। भटमामान आमकां आमगेले गुरुमठांतु जे मंत्राचे उपदेशु कर्मांग कशी कर का ते दिल्ली सूचनेप्रमाणे उपदेशाप्रमाणे सर्व कार्य करून आमी दिताचे म्हणून तुमकां आमगेले देवाचेर विश्वास दवरून आमी रामचंद्राचेर विश्वास दवरून तुमकां दिल्लेली जबाबदारी आतां तुमकां तेंचे फल तुमी दिल्लें फल तुमकां दिलें घेतलें न्ही तुमी हां तशें दवरून घेया तुमकां तें आतां यज्ञाचें फल दिवचें देवान। आज तुमी हांगा लघुविष्णू महाविधान म्हूण केलें। पवमान अत्यंत परमात्माक महाविष्णुक अत्यंत श्रेष्ठतम अनेक इमे मंत्राः मंगलमयाः पवमान मंत्राः कामदुघाः सुधास्यन्धिनश्च इमे मंत्राः ऐहिकामिष्मिकश्च सुखम अस्मभ्यं दिशतु। आमी देवा पांय पडो भितरी कष्ट दी म्हूण कोण्णे मागना मागतावे कोण्णे मागतले हात उगडा पुरव्या कोण्णे मागना देवाले पांय पडो भितर आमी खंयची म्हळ्यार म्हाका तें दी हें दी सूख दी आरोग्य दी कसल सांगचें म्हूण ना तें जाल्यार तें मागका जाल्यार आमी ताका तशी चलका देवाले अर्चनं वंदनं दास्यं सख्यम आत्मनिवेदनं तसल ती देवालेगी श्रद्धेन भक्तीन प्रीतिपूर्वक हो आमगेल घरा कडचे यजमान आमी कशी प्रितीन पळयता की तशी आमगेल देवाक बी तशींची प्रितीन पळयलें म्हणून जाल्यार तोच देवो इमे मंत्राः ऐहिकामुष्मिकांश्च इहदल्ली इहांतु आमकां आशिल्लें तेन्ना सुख परांत मोक्ष दिवता तसल देव एकू म्हळ्यार कोण आनी खंयचो देव न्हय काले विष्णु परमात्मा मात्र। तागेले पाप करचें पाप परिहार करचें बी तागेलें आसा पुण्य फल केलें ताजें फल बी दिवचें तागेलें गे आसा। हें दोन्ही कर्तव्य करचें आमकां मनुष्याक अमृत म्हणलें तेंच दिलें देवान ज्ञान तें आमी खंयची कर येता खंयची करचें ना म्हणलें तें ज्ञान आमकां दिवचें देखून आज तुमकां दिल्ली पूर्वजांनी तुमगेल महलगडेन केल्ली एक सेवेचें देव धर्म आचार विचार तें परिपालन करचें देखून आज हांगा हरिग्राम कसो म्हणटा हाका विष्णु लोकाचेर तुमी हांगा महाविष्णु केल्ले वर्जेलो हरिग्राम परमात्माल सन्निधी आसा। सीता अयोध्यापती रामचंद्र संगा वीरविठ्ठल म्हळ्यार कृष्ण परमात्मा द्वारका हांगा आसा। तसल द्वारके भितर आमगेले वसिष्ठ मुनी आमगेले गुरु आमकां। देवगुरु बृहस्पती आचार्य कशे आमगेल गुरुल उपस्थिती भितर तुमी हो यज्ञ करचे तुमकां मेळ्ळिलें हें अत्यंत पूर्वभावित तुमगेलें एक भाग्य हें। अस्सल हे मंत्रांतरी हवन केलें सर्व पाप विमोचन करता परमात्मा विष्णु। तस्सल हे 610 मंत्रान बाय अत्यंत खुशीचे मंत्र खंय ते। हे मंत्र म्हळ्यार देव निदन पडले जाल्यार तरी उठान बसता खंय। आमकां कशी मोबायलान पळत गेल्यार उठान बसता पळय चेडूं आनीक आमगेले विंगड तांगेले विंगड पळय देवाल कशी म्हणून पळया। हे मंत्र म्हळ्यारीची देव उठान राबता उठान बसता। कसल आयला कोण आयला मागीर भजक म्हणत खंय तसल ते भजकाक जाव कशील तसलें कसलें सुखम अस्मभ्यम दिशंतु आमकां सुख आरोग्य क्षेम हे दिवचे तसल देव कोण विष्णु परमात्मा। आमी वैष्णव केन्नाच विष्णू कसल यज्ञ तुमगेल्या हातान आज घडोवन घेतला म्हणून जाल्यार परमात्माक भारी संतृप्ती दिल्या। आनी हाज्यान करता आतां भटमामान तुमकां तुमी सकाळ दिल्लीच सुपार तुमकां दिल्या। प्रार्थना करून प्रसाद दित्त देव सुखम अस्मभ्यम ददंतु आमकां सर्वांक समाजाक सर्व तें सुख दिवत तसल देव महाविष्णू आमगेले भरशी उरनु आमकां कसन धन दिल्या तें धनाचो उपयोग असन सत्कर्म कोरनु आमगेले सुखाक कारण आरोग्याक जावका म्हणून जाल्यार उट्टू दुडू घेतल्यार आरोग्य मेळना। तांतून देवा थोडे दिवका तांतून एक थोडेशें देवाल कर्तव्य विनियोग केले रे आशिल धन खंयचें आसा आमगेले घरांत सुखाक आरोग्याक सर्व सन्मंगलाक कारण जाता। तसल यज्ञ तुमगेल्या हातान देवान घडोवन घेतला। परमपूज्य स्वाम्याल आशीर्वादू तुमकां मेळटा। हें प्रत्यक्ष दर्शन आनी तुमकां महाविष्णुलो देवाल प्रसाद मेळटा तितलें फल तुमकां तो देव अनुग्रह करता। देव बरें करता। उठान दाबा तुमगेल्या देवालय थंय प्रार्थना केल्लें आसा। आतां प्रार्थना करून प्रसाद दिता। पांय पडून रावा। ओम उद्यदादित्य संकाशं पीतवासदमच्युतं शङ्खचक्रगदापाणिं ध्यायेल् लक्ष्मीपतिं हरिं। दयानिधे भक्तवत्सला मुख्य प्राणांतर्गत महाविष्णु यज्ञनारायण तुगेल चरण सन्निधानांतु अशें हांगा स्थानीय सीतापती रामचंद्र वीरविठ्ठल मुख्य प्राण समस्त देवाले स्मरण कोरनु परमपूज्य स्वाम्याले अनुज्ञा घेवन तुज्या चरण सन्निधानांत आयज दिवसा समस्त गौडसारस्वत ब्रह्मवृंद मुंबई महानगरांतुले कर्नाटकांतुले गोमांतकांतुले अनेक कडच्यान आयल तसले आमगेले मठाचे शिष्यवृंद सर्व मेळून तुज्या चरण सन्निधींत आयज दिवसांतू प्रार्थना करून घेतात। हें पनवेल ग्रामा भितरे हरिग्राम म्हणले नामाभिधानान शांतिकुंज सेवाश्रम म्हणल्यार स्थापन जालो। तांतू विद्याधिराज चॅरिटेबल ट्रस्ट हें स्थापन जावन बी 25 वर्सां म्हणा फुडें आमकां केन्ना कसं रजत महोत्सव एक संस्कृत शब्द हो एक रजत महोत्सवाचो संदर्भ हे संदर्भाचेर हांगा परमपूज्य विद्याधीश स्वाम्यालें बी एक आगमन जालें। कित्याक म्हणल्यार पक्षा म्हालगड स्वाम्याले एक हांगाचे एक इच्छेचेर म्हळ्यार हांगा एक चातुर्मास कर का म्हणून तांगेले मनांत आशिल्लें तसले विचाराक परमपूज्य विद्याधीश स्वाम्याने गुरुल एक इच्छा परिपूर्ण कर का म्हणले उद्देशान अवनु वर्षाक हांगा चातुर्मासो सर्वांक एक समाज वृंदाक आदेश दिवन हांग चातुर्मासो तांगेले समाजात विनंती प्रमाण हांग निश्चित केलो। हे संयुक्तिक जावन एक रजत महोत्सवूय बी घडलो आनीक आकस्मिक जावन चातुर्मासो बी घडलो हांगा। असल एक योगायोगान हे दोन तरेचे हरिगुरु हरिग्राम म्हळ्यार हरिगुरु सेव करता तसले एक हे पुण्यतम क्षेत्र जावन परिवर्तन जालें। हे संदर्भाचेर काही एक धार्मिक विधिविधान कोरका अशें म्हणलें एक संकल्प परमात्मा वीरविठ्ठलालो संकल्प तशें स्वाम्यांक बी एक तूं प्रेरण दिवन समाजाचे बी हें एक करचे बद्दल बी एक सर्व पूर्व तयार करून आज दिवसा आज तिसरे दिवसाक हें महाविष्णू जप होम विधान तुगेल्या सन्निधानान समर्पण करचे बद्दल सकाळी बी आम देवा लागीं 11 यजमान 11 कुंडा 11 होम कुंडाक 11 यजमान जावन 11 यजमानांनी तांगेल्या कुटुंबात बरेपणा बद्दल आयच्या दिवसा तुगे सन्निधींतू लघु विष्णू जप होम करचे बद्दल संकल्प केलो। परमात्माला प्रार्थना करून गुरुला आशीर्वाद घेवन हांगा आराम केलो तसं कर्तव्य परिपूर्णता पर्यंत अत्यंत सुनिश्चित योग्य रीतीन हे यजमानांक योग्य रीतीन तूं बुद्धी प्रेरणा दिवन घेवन ब्राह्मण पुरस्सर जावन तुगे सन्निधीन सर्व सेवा अर्पण करून घेतली असेल देवा। जाल्यार कर्मणा मनसा वाचा काया वाचा मनसा हे यज्ञ कर्मांतू पूजा कर्मांतू खंयचेच एक यजमान सहित ब्राह्मण द्वारा कायिक वाचिक मानसिक ज्ञानान अज्ञानान प्रमादान तुगेले पूजा विधानांत म्हूण जावं हवन विधानांत म्हूण जावं कसले आमगेले निमित्यान लोक लोप दोश घडील आसले तरीची सर्व तूं अपराध क्षम करका देवा। अनेक यजमानान हांगा तांगेले कुटुंबात बऱ्यापणा बद्दल एक व्हड शुभ अवसर मेळ्ळा आमकां। परमपूज्य स्वाम्याल आगमन जालें आनी देवाली रामदेवा आली आनी वीर विठ्ठल सन्निधेचो हो श्रावण मासो अत्यंत खंयचेंच यज्ञ कर्म आरंभ करचेक अथवा खंयचे व्रत व्रतादी आरंभ करचेक श्रावण मासो श्रेष्ठ सांगितलं आसा। तस्सली हे प्रथम दिवस धरून आज तिसरे दिवसाक आज महाविष्णू विधान तुझ्या सन्निधानान सर्व यजमानाने तुझ्या सन्निधानान समर्पण केले जल देवा केलेली विधिविधानात कसली चूक जाल तरी तूं क्षम करून तुला सोन दिवका। जगदेक पितृमात्र गती ही आमकां आमगेल्या घरा कडेन आम बाप आसलो तरीचे तूं आमकां सर्वांक जगत पिता तूंचे आमकां सर्वतरेन धन धान्य आरोग्य दितल तसल देव तुगेल प्रित्यर्थ आज केल्ली तसल हे महाविष्णू म्हळ्यार पवमानांचे पारायण पूर्वक अधिक मासान तूं पारायण आरंभ जाल्लें परत आनी आज थोड पारायण आरंभ करून तुगे सन्निधानांत हे प्रत्येक मनशान हांगा यजमानाने लघुविष्णू विधान समर्पण केल्लें आसा। हज्जन करता तुगेल्या सन्निधानांत अनेक यजमानांनी तांकां तांगेले मनोरथ सिद्धी जावचे बद्दल केलेली यज्ञान आनी तुका अत्यंत प्रीतिकर आनी अत्यंत संतुष्टदायक जावन आशिल्लें तसलें हे एतत् पुण्यं पापहरं रोगं मृत्यु भयापहं पठतां शृण्वतां चैव ददाति परमांगतिं पवमान कल्पान सांगिल्ले प्रमाणे हे मंत्र कोण म्हणता अथवा कोण हे अध्ययन उद्घोष करता कोण ऐकता कोण श्रवण करता कोण हे अभित्सुमुखांतर आपणाले यज्ञमुखांतर मगेले हे एक यज्ञकुंडा भितर आपणाले पुन्हा मंत्रान हे हवन करतके हवनात इष्टसिद्धिदम सर्वत्रेच आपण तांगेले कसन तांगेले मनान तुली इच्छा आसा ते भक्ताले इच्छे परिपूर्ण करता म्हणले तुगेले एक पवमान कल्पान तूं सांगिल्लें आसा। म्हणा फुडें तेचे फलाचे अपेक्षित दवरगेन आमगेले मनुष्य बुद्धी तसली कितकी म्हळ्यार रे आमकां तूं तर तुगेले येद्रार आपूण म्हणून जाल्यार आमी खंयची मागची आसा ते आमकां गोत्त उरना जाल्यार ही मनुष्याले एक अज्ञान आशिल्ल्या वेल्यान आमकां आमगेली इच्छा आमगेली आशा चड आशिल्ल्या वेल्यान तुगे सन्निधानांत अनेक यजमानांनी तुगे सन्निधींतो केलेली यज्ञ हो परिपूर्ण रितीर तूं स्वीकार करूं एका देवा तुगेले अनुग्रहान कुटुंबान तांग तांगेले इह जन्माचे जन्म जन्मांतरां केलेले सर्व पाप तूं परिहार कर का देवा। मुंबयंत उरतात अनेक कडेन आहे आयज पुरा यजमान मुंबयंत उरतले गोवा उरतले सयत म्हणा फुडें तांग तांगेले कर्तव्य क्षेत्रां भितर जे तांग तांग कसले न्यूनता आसा ही तुगेले अनुग्रहान करता सर्व ती न्यूनता परिहार करून चलो वचून दिवन सर्व तांगेले उद्योग व्यवहार वृत्ती क्षेत्र अथवा वैदिक वृत्ती करतले सयत पौरोहित्य करतले सयत पौरोहित्य करतल्यांक बी जालें तरी तांकां एक देवपूजा नित्य निरंतर नित्यानुष्ठान करून तर यजमान वर्गा वचून तांणी केलेले कर्तव्यान यजमानाक बी समाधान जावका जेना तांगेले देवार उडगास करून दिलेले आशीर्वादान यजमान वृद्धाक भ्रंज बरी घडका आनी ते निमित्तान ते यजमान वृंदालो पुरोहित संबंधो बरे रितीन चलोसून दिवका। गोमांतकान सान बी आयिल्ले सयत तांणी बी यजमानत्व स्वीकार केलें तांगेले कुटुंबांत कसले दुरारिश्टांतले परिहार जावन सर्व यजमानांक 11 यजमानाले 11 स्थानांचे तांकां ग्रह कसले ग्रहांची पूर्ण प्रसन्नता प्राप्त जावन सर्वांक आयुष्य आरोग्य सुख सौभाग्य प्राप्त कर अशींच आमगेलो संस्थान गोकर्ण पर्तगाळी जीवोत्तम मठ आमगेले एक गुरु परंपरा तो संबंधो आमगेले आत्म पिळीगेन पर्यंत अशी आमगेले देव आमगेले गुरु आमगेले स्वामी आमगेले म्हालगडे म्हणली ही सद्भावना संघटना तांचे एक परिचय ताचे संबंधो बरे रितीन दवरून घेवन मुखावेल पिळगेक आमगेले भारत देशान जन्म आयिल्ले एक हाजे एक सार्थक्य जीवन चलोवन व्हरतसले संदर्भ दैवता सानिध्य तुगेले अनुग्रहान प्राप्त जावन जावका आनीक परमपूज्य स्वाम्यांक उत्तम तरे आरोग्य मुखार तांगेले नियोजित सर्व कर्तव्यां भितरे उत्तरोत्तर यश तुगेले अनुग्रहान घडोवन दिवन तांकां बी सर्व तांगेले मनोभिमान तांगेले एक विजय कर्तव्यां भितर प्राप्त करून चलोसून दिवका अशी मठाचो सामयालो संबंधो आमगेले समाजान बरे रितीन दवरून घेवन सर्व तरे संसारान तुजले सर्व क्लेश परिहार करून घेवचे गुरु मुखांतर मार्गदर्शन घेवन तांगेले जीवनान तांकां सुख मेळत तशें अनुग्रह कर देवा। फाल्यां दिवसान तूं राम तारक मंत्राचे हवन आसा तेवीन जालें तरी 3 दिवस पर्यंत प्रत्येक यजमान अत्यंत तृप्त जावन गेल्लो आसा तेच प्रमाणाचेर फाल्यां दिवसाकय अनेक यजमान आसाय तांगेले बी म्हणून सिद्धी करून फाल्यां अयोध्या निर्माण जाता हांगा रामतारक यज्ञांचे हवन फाल्यां बरे रितीन जावन सर्व हे 4 दिवसा यज्ञांचे पूर्ण श्रेय आमगेल्या समाजाक प्राप्त कर सर्वारक्षण कर सर्वांक उद्धार करून बरेपण करून चलो सुंदी देवा। महाविष्णू अनुग्रह कर रक्षण कर बरे कर। मनसा चिंतितं कार्यं चिंतिताश्च मनोरथाः देवद्विज प्रसादेन सर्वे अर्था भवन्तु ते सत्याः सन्तु यजमानस्य कामाः। आचार्यः आवाहित देवतानां पंचोपचार प्रसन्न पूजनं च करिष्ये। उद्यदादित्य संकाशं पीतवासतमच्युतं शंखचक्रगदापाणिं ध्यायेल्लक्ष्मीपतिं हरिं। श्रीमहाविष्णवे नमः। ध्यायामि गन्धं समर्पयामि, पत्रं समर्पयामि, पुष्पं समर्पयामि, धूपं समर्पयामि, दीपं नैवेद्यं ताम्बूलं नीराजनं मन्त्रपुष्पाञ्जलिं समर्पयामि। प्रसन्न पूजनेन भगवान् महाविष्णुप्रियतां कृष्णार्पणमस्तु। ओम भूः आ शालिग्राम गण सकल दवरा। ओम यान्तु देवगणाः सर्वे पूजामादाय पार्थिवीम् इष्टकाम प्रसिद्ध्यर्थं पुनरागमनाय च आवाहित महाविष्णुं विसर्जयामि। मुञ्चन्त्वसः फलेन फलितं सर्वं त्रैलोक्यं सचराचरो तस्मात् फलप्रदानेन सफलाश्च मनोरथाः। ॐ सहि रत्नानि दाशुगे स्वाति सविता भगाः तं भागं चित्रमीमहे। ॐ श्रिये जातश्रिय आन्द्रियाय श्रियं वयोजरितृभ्यो ददाति श्रियं वसानामृतत्वमायन् भवन्ति सत्याः समिथामि तद्रौ। ॐ दीर्घतमामते योजुजुर्वान्दशमे युगे अपामर्थं यतीनां ब्रह्मा भवति सारथिः। कालच्या वारी नम्र प्रकारे या यजमानी कापून घ्या। घेऊ ना। विद्याधिराजतीर्थानां स्तोत्रं सम्पत्प्रदायकं विनिर्मितं गिरीशेन मध्वमाधवभक्तिदम्। वेदवेदान्ततर्कादि शास्त्रज्ञो यो निरोधनः तं श्रीमदिन्दिराकान्ततीर्थं। वन्दे तपोनिधिम्। ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ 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 ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ, ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಶ್ರೀಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ, ಶ್ರೀಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ, ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ, ಹರಿ ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ, ಭಕ್ತಿಯಿರಬೇಕು ಜ್ಞಾನಪೂರ್ವಕ ಮುಕ್ತಿಯೇ ನಿಜ ಸುಖವೆಂಬೀ ತತ್ವವ ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ, ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ, ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ, ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ, ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ, ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ, ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ, ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ, ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ, ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ, ವಂದಿಸಿರೋ ವಂದಿಸಿರೋ. स्वामी महाराज की जय। जीवोत्तम मठाधीश की जय। हा ट्रायपॉडला लावून दे समोर। हॅलो जीवोत्तम तीर्थांक गोचरो जाल्लो शिलानदे तटांतो यतिवर्यांक सेवे घेवच्याक यतिवर्यांक सेवे घेवच्याक परतदाळी तुरबलो श्री हरी वीर विठ्ठला परतगाळी वीर विठ्ठला वीर विठ्ठला परतगाळी वीर विठ्ठला कुंडलीक प्रिय पावन मूर्ती पांचजन्य धरो पांडव पक्षु वीर विठ्ठला परतगाळी वीर विठ्ठला वीर विठ्ठला विठ्ठला विठ्ठला। विद्याधिराजतीर्थानां करकञ्जसमुद्भवम् विद्याधीश गुरुं वन्दे मधुविद्या प्रवृद्धये मधुविद्या प्रवृद्धये। विद्याधिराज बुद्धि अविद्याधीशा नमो नमो ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ। ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿ। ಪೀಠದಿ ಮೇರೆವಾ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೇರೆವಾ ದಿವ್ಯ ಗುರುಗಳ ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ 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 ನಮೋ. ವಿದ್ಯಾಧಿರಾಜರ ಕರದಿಂದ ಕುಶಾವತಿ ನದಿ ತೀರದಲ್ಲಿ ಉದಯವಾದ ಜ್ಞಾನದ ಕಡಲು ವಿದ್ಯಾಧೀಶರ ಪಾದ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ ಗುರುವರಿಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಬಂದ ಕಡೆಯೋ ಇಂದಿರಾ ಕಾಂತ ಕಾಮಿತ ಪದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ಗೊರಕಾನಾಥ ಚಿತ್ತಿಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಪರಮ ಪಾವನ ದರುಶನದಿಂದ ಪರಮ ಪಾವನ ದರುಶನದಿಂದ ಕಾಯಲೆಮ್ಮನು ಅನವರತ ಕಾಯಲೆಮ್ಮನು ಅನವರತ. ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ವಿದ್ಯಾಧೀಶರ ದಿವ್ಯ ಚರಣಕ್ಕೆ ನಮೋ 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 ನಮೋ. ರಾಮ ವಿಠಲ ಪಾದ ಕಮಲದಿ ರಂಗನಂದದಿ ಸದಾ ನಿರತ ಶಮದಮಾದಿಗಳ ಸಾಧನದಿಂದ ರಮಾವಲ್ಲಭನ ಭಕ್ತಿ ಪೂರ್ಣರ ನಮೋ ನಮೋ ಗುರುವರಿಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಬಂದ ಕಡೆಯೋ ಇಂದಿರಾ ಕಾಂತ ಕಾಮಿತ ಪ್ರದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ. ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ವೈರಾಗ್ಯ ನಿಧಿಯ ಪರಮಹಂಸರ ಆ ಹರಿಯ ಮಹಿಮೆಯ ತಿಳಿಸಲೆಂದು ಸಕಲ ಸಜ್ಜನರ ಸಲಹಿರೆಂದು ವಿಷ್ಣುದಾಸನು ಶರಣೆಂದು ಮಣಿದನು ಹರಿಗುರು ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ ಗುರುವರಿಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಗುರುವರಿಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ನಿಮ್ಮ ಪಾದದ ದರುಶನದಿಂದ ನಿಮ್ಮ ಪಾದದ ದರುಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ ಬಂದ ಕಡೆಯೋ ಇಂದಿರಾ ಕಾಂತ ಕಾಮಿತ ಪ್ರದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಬಂದ ಕಡೆಯೋ ಇಂದಿರಾ ಕಾಂತ ಕಾಮಿತ ಪ್ರದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. Thank you. गोकर्ण मठाधीश पर्तगाणी जीवोत्तम तीर्थ द्वारकनाथा तीर्थ विद्याधिराज तीर्थ। जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश। पद्मनाभाले शिष्य इंदिरा तीर्थ महामुनिवर श्री कमलनाथ तीर्थ पद्मनाभाले शिष्य इंदिरा तीर्थ महामुनिवर श्री कमलनाथ तीर्थ कमलनाथाले शिष्य द्वारका तीर्थ द्वारकनाथांगेले विद्याधिराज तीर्थ। जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश। कांताले ग्रंथ भारी सुंदर द्वैत मंडन आणि द्वैतार्थ मंजरी इंदिरा कांताले ग्रंथ भारी सुंदर द्वैत मंडन आणि द्वैतार्थ मंजरी संस्कृत साहित्य उत्तम पंडिता संस्कृत साहित्य उत्तम पंडिता शिष्य जनांगेले प्रेम अखंडित शिष्य जनांगेले प्रेम अखंडित। जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश। पर्तगाळी कुशामती नैचेते तीरांतु रघुरामचंद्रु श्री विठ्ठलु मठांतु पर्तगाळी कुशामती नैचेते तीरांतु रघुरामचंद्रु श्री विठ्ठलु मठांतु विद्याधिराजाले नित्य पूजनेतु संत श्रीनिवासु सारस्वत उन्नतींतु। जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश पर्तगाळी जीवोत्तम तीर्थ द्वारकनाथा तीर्थ विद्याधिराज तीर्थ। जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश। विद्याधिराज प्रपत्तिः। विद्याधिनाथं विजयाख्यरामं श्रीविठ्ठलं वीरमनाथनाथं कायेन वाचा मनसा भजन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। वेदान्तसच्छास्त्रपुराणनिष्ठं वेदान्तिनं रामपदाब्जभृङ्गं कारुण्यपूर्णं निजधर्मयुक्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। श्रीराघवेन्द्रं परितोषयन्तं श्रीशप्रियं सद्गुणशीलवन्तं तं पर्तगाळि सुयतिं गुणाढ्यं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। भूक्रोडभक्तं गुरुपुङ्गवन्तं स्मेराननं निर्मलशुद्धगात्रं विद्यार्थिसंसेयपदारविन्दं तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। श्रीरामनामामृतलेखयज्ञं गौडाख्यसारस्वतविप्रवर्यैः कृतं तु यत्प्रेरणया पवित्रं तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। गंगोत्री दामोदर कुण्डयात्रा भक्त्या कृतायेन मुकुन्द प्रीत्यै गंगोद्भवाङ्घ्रिं सततं नमन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। जीवोत्तमो योऽभिनवेति वित्तः ज्योतिष्यतन्त्रागमकोविदश्च जीवोत्तमानन्दकुलोद्वहन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। श्रीकृष्ण नारायण वासुदेवं सम्पूर्णप्रज्ञं परिपूजयन्तं श्रीद्वारकानाथकराब्जजातं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। विद्याधिराजतीर्थानां स्तोत्रं सम्पत्प्रदायकं विनिर्मितं गिरीशेन मध्वमाधवभक्तिदम्। ವೇದ ವೇದಾಂತ ತರ್ಕಾದಿ ಶಾಸ್ತ್ರಜ್ಞೋ ಯೋ ನಿರೋಧನಃ ತಂ ಶ್ರೀಮದಿಂದಿರಾಕಾಂತತೀರ್ಥಂ ವಂದೇ ತಪೋನಿಧಿಂ. ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ, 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 ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ, ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ, ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ, ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ, ಹರಿ ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ, ಭಕ್ತಿ ಇರಬೇಕು ಜ್ಞಾನಪೂರ್ವಕ ಮುಕ್ತಿಯೇ ನಿಜ ಸುಖವೆಂಬೀ ತತ್ವವ ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ, ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ, ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ, ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ, ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ, ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ, ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ, ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ, ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ, ವಂದಿಸಿರೋ ಯತಿವರರ, ಹಸಿರೋ ಯತಿವರರ ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ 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 ಯತಿವರರ ವಂದಿಸಿರೋ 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 ಯತಿವರರ. ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ ಪಾಂಚಜನ್ಯಧರು ಪಾಂಡವ ಪಕ್ಷು ವೀರ ವಿಠಲ ಪತಗಾಳಿ ವೀರ ವಿಠಲ ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ. विश्वव्यापको है विश्वाचे विप्रांक प्रियो विश्वव्यापको है विश्वाचे विप्रांक प्रियो विश्वकारणो विश्वरूपाधरो विश्वकारणो विश्वरूपाधरो विश्वनाथ प्रियो विश्वंभरु हरि वीर विठ्ठला ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ ಪಾಂಚಜನ್ಯಧರು ಪಾಂಡವ ಪಕ್ಷು ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ. भारी दयाळो करता भाविकांक सांभाळो शोक नाशको भारी दयाळो करता भाविकांक सांभाळो शोक नाशको तू सुखदायक भक्तांक सोणा तू सुखदायक भक्तांक सोणा दीनांचो नाथ श्री विठ्ठलो वीर विठ्ठला ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ ಪಾಂಚಜನ್ಯಧರು ಪಾಂಡವ ಪಕ್ಷು ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ. जीवोत्तम तीर्थांक गोचरु जल्लो शिलानरे तटांतो जीवोत्तम तीर्थांक गोचरु जल्लो शिलानरे तटांतो यतिवर्यांक सेवे घेवचाक यतिवर्यांक सेवे घेवचाक ಪರ್ತಗಾಳಿ ತುರಬ್ಲೋ ಶ್ರೀಹರಿ ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ. पांचजन्य धरू पांडव पक्षु वीर विठ्ठला पर्तगाळी वीर विठ्ठला वीर विठ्ठला विठ्ठला विठ्ठला। विद्याधिराजतीर्थानां करकञ्जसमुद्भवम् विद्याधीश गुरुं वन्दे मधुविद्या प्रवृद्धये मधुविद्या प्रवृद्धये। कमलानाथ दारितोर द्वारकानाथ विद्येय विद्याधिराज बुद्धिय विद्याधीशा। नमो नमो ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ। ಬಂದ ಕಡೆಯೋ ಇಂದಿರಾಕಾಂತ ಕಾಮಿತ ಫಲ ಕಮಲಾನಾಥ ದಾರಿತೋರ ದ್ವಾರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ। ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೆರೆವ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೆರೆವ ದಿವ್ಯ ಗುರುಗಳ ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ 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 ನಮೋ। ವಿದ್ಯಾಧಿರಾಜರ ಕರದಿಂದ ಕುಶಾವತಿ ನದಿ ತೀರದಲ್ಲಿ ಉದಯವಾದ ಜ್ಞಾನದ ಕಡಲು ವಿದ್ಯಾಧೀಶರ ಪಾದ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ। ಬಂದ ಕಡೆಯೋ ಇಂದಿರಾಕಾಂತ ಕಾಮಿತ ಫಲ ಕಮಲಾನಾಥ ದಾರಿತೋರ ದ್ವಾರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ। ಪರಮ ಪಾವನ ದರ್ಶನದಿಂದ ಪರಮ ಪಾವನ ದರ್ಶನದಿಂದ ಕಾಯಲೆಮ್ಮನು ಅನವರತ ಕಾಯಲೆಮ್ಮನು ಅನವರತ ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ವಿದ್ಯಾಧೀಶರ ದಿವ್ಯ ಚರಣಕ್ಕೆ ನಮೋ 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 ನಮೋ। ರಾಮ ವಿಠಲ ಪಾದ ಕಮಲದಿ ರಂಗನಂದದಿ ಸದಾ ನಿರತ ಶಮದಮಾದಿಗಳ ಸಾಧನದಿಂದ ರಮಾವಲ್ಲಭನ ಭಕ್ತಿ ಪೂರ್ಣರ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ। ಪಾರ ಒಡೆಯರಿಗೆ. ಬಂದ ಕಳೆಯೋ ಇಂದಿರಾ ಕಾಂತ ಕಾಮಿತ ಪ್ರದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ವೈರಾಗ್ಯ ನಿಧಿಯ ಪರಮಹಂಸರಾ. ಆ ಹರಿಯ ಮಹಿಮೆಯ ತಿಳಿಸಲೆಂದು ಸಕಲ ಸಜ್ಜನರ ಸಲಹಿರೆಂದು ವಿಷ್ಣುದಾಸನು ಶರಣೆಂದು ಮಣಿದನು ಹರಿಗುರು ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ ಗುರುವರಿಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಗುರುವರಿಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ. ಬಂದ ಕಳೆಯೋ ಇಂದಿರಾ ಕಾಂತ ಕಾಮಿತ ಪ್ರದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಬಂದ ಕಳೆಯೋ ಇಂದಿರಾ ಕಾಂತ ಕಾಮಿತ ಪ್ರದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಪರ್ತಗಾಳಿ ಜೀವೋತ್ತಮ ತೀರ್ಥ ದ್ವಾರಕನಾಥ ತೀರ್ಥ ವಿದ್ಯಾಧಿರಾಜ ತೀರ್ಥ. ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ. ಪದ್ಮನಾಭಾಲೆ ಶಿಷ್ಯ ಇಂದಿರಾ ತೀರ್ಥ ಮಹಾಮುನಿವರ ಶ್ರೀ ಕಮಲನಾಥ ತೀರ್ಥ ಪದ್ಮನಾಭಾಲೆ ಶಿಷ್ಯ ಇಂದಿರಾ ತೀರ್ಥ ಮಹಾಮುನಿವರ ಶ್ರೀ ಕಮಲನಾಥ ತೀರ್ಥ ಕಮಲನಾಥಾಲೆ ಶಿಷ್ಯ ದ್ವಾರಕಾ ತೀರ್ಥ ದ್ವಾರಕನಾಥಾಂಗೆಲೆ ವಿದ್ಯಾಧಿರಾಜ ತೀರ್ಥ. ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ. ಇಂದಿರಾ ಕಾಂತಾಲೆ ಗ್ರಂಥ ಬಾರಿ ಸುಂದರ ದ್ವೈತ ಮಂಡನ ಆನಿ ದ್ವೈತಾರ್ಥ ಮಂಜರಿ ಇಂದಿರಾ ಕಾಂತಾಲೆ ಗ್ರಂಥ ಬಾರಿ ಸುಂದರ ದ್ವೈತ ಮಂಡನ ಆನಿ ದ್ವೈತಾರ್ಥ ಮಂಜರಿ ಸಂಸ್ಕೃತ ಸಾಹಿತ್ಯ ಉತ್ತಮ ಪಂಡಿತ ಸಂಸ್ಕೃತ ಸಾಹಿತ್ಯ ಉತ್ತಮ ಪಂಡಿತ ಶಿಷ್ಯ ಜನಾಂಗೆಲೆ ಪ್ರೇಮ ಅಖಂಡಿತ ಶಿಷ್ಯ ಜನಾಂಗೆಲೆ ಪ್ರೇಮ ಅಖಂಡಿತ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ. ಪರ್ತಗಾಳಿ ಕುಶಾಮತಿ ನೈಚತೆ ತೀರಾಂತು ರಘುರಾಮಚಂದ್ರು ಶ್ರೀ ವಿಠಲು ಮಠಾಂತು ಪರ್ತಗಾಳಿ ಕುಶಾಮತಿ ನೈಚತೆ ತೀರಾಂತು ರಘುರಾಮಚಂದ್ರು ಶ್ರೀ ವಿಠಲು ಮಠಾಂತು ವಿದ್ಯಾಧಿರಾಜಾಲೆ ನಿತ್ಯ ಪೂಜನೇತು ಸಂತ ಶ್ರೀನಿವಾಸು ಸಾರಸ್ವತ ಉನ್ನತೀಂತು ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಪರ್ತಗಾಳಿ ಜೀವೋತ್ತಮ ತೀರ್ಥ ದ್ವಾರಕನಾಥ ತೀರ್ಥ ವಿದ್ಯಾಧಿರಾಜ ತೀರ್ಥ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ. विद्याधिराज प्रपत्तिः। विद्याधिनाथं विजयाख्यरामं श्रीविठ्ठलं वीरमनाथनाथं कायेन वाचा मनसा भजन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। वेदान्त सच्छास्त्र पुराणनिष्ठं वेदान्तिनं रामपदाब्जभृङ्गं कारुण्यपूर्णं निजधर्मयुक्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। श्रीराघवेन्द्रं परितोषयन्तं श्रीशप्रियं सद्गुणशीलवन्तं तं पर्तगाळि सुयतिं गुणाढ्यं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। भूक्रोडभक्तं गुरुपुङ्गवन्तं स्मेराननं निर्मलशुद्धगात्रं विद्यार्थिसंसेयपदारविन्दं तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। श्रीरामनामामृतलेखयज्ञं गौडाख्यसारस्वतविप्रवर्यैः कृतं तु यत्प्रेरणया पवित्रं तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। गंगोत्री दामोदर कुण्डयात्रा भक्त्या कृता येन मुकुन्द प्रीत्यै गंगोद्भवाङ्घ्रिं सततं नमन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। जीवोत्तमो योऽभिनवेति वित्तः ज्योतिष्यतन्त्रागमकोविदश्च जीवोत्तमानन्दकुलोद्वहन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। श्रीकृष्ण नारायण वासुदेवं सम्पूर्णप्रज्ञं परिपूजयन्तं श्रीद्वारकानाथकराब्जजातं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। विद्याधिराजतीर्थानां स्तोत्रं सम्पत्प्रदायकं विनिर्मितं गिरीशेन मध्वमाधवभक्तिदम्। वेद वेदान्त तर्कादि शास्त्रज्ञो यो निरोधनः तं श्रीमदिन्दिराकान्ततीर्थं वन्दे तपोनिधिम्। ವಂದಿಸಿರೋ ಯತಿವರರ ವಂದಿಸಿರೋ ಯತಿವರರ ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ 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 ಯತಿವರರ ವಂದಿಸಿರೋ ಯತಿವರರ. ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನ. ಎನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ. ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ. ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ, ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಹರಿ ಸರ್ವೋತ್ತಮ ವಾಯು ಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ. ಹರಿ ಸರ್ವೋತ್ತಮ ವಾಯು ಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ. ಭಕ್ತಿ ಇರಬೇಕು ಜ್ಞಾನಪೂರ್ವಕ ಮುಕ್ತಿಯೇ ನಿಜ ಸುಖವೆಂಬೀ ತತ್ವವ ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ, ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ, ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ. ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ. ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ, ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ, ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ, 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 ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ, ವಂದಿಸಿರೋ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ, ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ, ಪಾಂಚಜನ್ಯಧರು ಪಾಂಡವ ಪಕ್ಷು ವೀರ ವಿಠಲ ಪತಗಾಳಿ, ವೀರ ವಿಠಲ, ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ, ವೀರ ವಿಠಲ. विश्वव्यापको है विश्वाचे विप्रांक प्रियो। विश्वव्यापको है विश्वाचे विप्रांक प्रियो। विश्वकारणो विश्वरूपाधरो। विश्वकारणो विश्वरूपाधरो। विश्वनाथ प्रियो विश्वंभरु हरि वीर विठ्ठला पर्तगाळि वीर विठ्ठला। कुंडलीक प्रिय पावन मूर्ति पांचजन्यधरु पांडव पक्षु वीर विठ्ठला पर्तगाळि वीर विठ्ठला। करता भाविकांक सांभाळो शोक नाशको। भारी दयाळो करता भाविकांक सांभाळो शोक नाशको। तू सुखदायक भक्तांक सोणा। तू सुखदायक भक्तांक सोणा। दीनांचो नाथ श्री विठ्ठलो वीर विठ्ठला पर्तगाळि वीर विठ्ठला। कुंडलीक प्रिय पावन मूर्ति पांचजन्यधरु पांडव पक्षु वीर विठ्ठला पर्तगाळि वीर विठ्ठला। तीर्थांक गोचरु जल्लो शिलान रे तटांतो। जीवोत्तम तीर्थांक गोचरु जल्लो शिलान रे तटांतो। यतिवर्यांक सेवे घेवचाक। यतिवर्यांक सेवे घेवचाक। पर्तगाळी तुरापलो श्री हरी वीर विठ्ठला पर्तगाळी वीर विठ्ठला। वीर विठ्ठला पर्तगाळी वीर विठ्ठला। कुंडलीक प्रिय पावन मूर्ति पांचजन्यधरु पांडव पक्षु वीर विठ्ठला पर्तगाळि वीर विठ्ठला। वीर विठ्ठला विठ्ठला विठ्ठला। विद्याधिराजतीर्थानां करकञ्जसमुद्भवम् विद्याधीश गुरुं वन्दे मधुविद्या प्रवृद्धये मधुविद्या प्रवृद्धये। विद्याधिराज बुद्धिय विद्याधीश। नमो नमो ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ. ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೆರೆವ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೆರೆವ ದಿವ್ಯ ಗುರುಗಳ ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ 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 ನಮೋ. ವಿದ್ಯಾಧಿರಾಜರ ಕರದಿಂದ ಕುಶಾವತಿ ನದಿ ತೀರದಲ್ಲಿ ಉದಯವಾದ ಜ್ಞಾನದ ಕಡಲು ವಿದ್ಯಾಧೀಶರ ಪಾದ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಬಂದ ಕಳೆಯೋ ಇಂದಿರಾಕಾಂತ ಕಾಮಿತ ಪದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ಗೊರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಪರಮ ಪಾವನ ದರ್ಶನದಿಂದ ಪರಮ ಪಾವನ ದರ್ಶನದಿಂದ ಕಾಯಲೆಮ್ಮನು ಅನವರತ ಕಾಯಲೆಮ್ಮನು ಅನವರತ ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ವಿದ್ಯಾಧೀಶರ ದಿವ್ಯ ಚರಣಕ್ಕೆ ನಮೋ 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 ನಮೋ. ರಾಮ ವಿಠಲ ಪಾದ ಕಮಲದಿ ರಂಗನಂದದಿ ಸದಾ ನಿರತ ಶಮದಮಾದಿಗಳ ಸಾಧನದಿಂದ ರಮಾವಲ್ಲಭನ ಭಕ್ತಿ ಪೂರ್ಣರ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಬಂದ ಕಳೆಯೋ ಇಂದಿರಾಕಾಂತ ಕಾಮಿತ ಪ್ರದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದೊರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ವೈರಾಗ್ಯ ನಿಧಿಯ ಪರಮಹಂಸರ ಆ ಹರಿಯ ಮಹಿಮೆಯ ತಿಳಿಸಲೆಂದು ಸಕಲ ಸಜ್ಜನರ ಸಲಹಿದೆಂದು ವಿಷ್ಣುದಾಸನು ಶರಣೆಂದು ಮಣಿದನು ಹರಿಗುರು ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ ಬಂದ ಕಳೆಯೋ ಇಂದಿರಾಕಾಂತ ಕಾಮಿತ ಪ್ರದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ ಬಂದ ಕಳೆಯೋ ಇಂದಿರಾಕಾಂತ ಕಾಮಿತ ಪ್ರದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಪರ್ತಗಾಣಿ ಜೀವೋತ್ತಮ ತೀರ್ಥ ದ್ವಾರಕನಾಥ ತೀರ್ಥ ವಿದ್ಯಾಧಿರಾಜ ತೀರ್ಥ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ. ಪದ್ಮನಾಭಾಲೆ ಶಿಷ್ಯ ಇಂದಿರಾ ತೀರ್ಥ ಮಹಾಮುನಿವರ ಶ್ರೀ ಕಮಲನಾಥ ತೀರ್ಥ ಪದ್ಮನಾಭಾಲೆ ಶಿಷ್ಯ ಇಂದಿರಾ ತೀರ್ಥ ಮಹಾಮುನಿವರ ಶ್ರೀ ಕಮಲನಾಥ ತೀರ್ಥ ಕಮಲನಾಥಾಲೆ ಶಿಷ್ಯ ದ್ವಾರಕಾ ತೀರ್ಥ ದ್ವಾರಕನಾಥಾಂಗೆಲೆ ವಿದ್ಯಾಧಿರಾಜ ತೀರ್ಥ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ. ಇಂದಿರಾಕಾಂತಾಲೆ ಗ್ರಂಥ ಬಾರಿ ಸುಂದರ ದ್ವೈತ ಮಂಡನ ಆನಿ ದ್ವೈತಾರ್ಥ ಮಂಜರಿ ಇಂದಿರಾಕಾಂತಾಲೆ ಗ್ರಂಥ ಬಾರಿ ಸುಂದರ ದ್ವೈತ ಮಂಡನ ಆನಿ ದ್ವೈತಾರ್ಥ ಮಂಜರಿ ಸಂಸ್ಕೃತ ಸಾಹಿತ್ಯ ಉತ್ತಮ ಪಂಡಿತ ಸಂಸ್ಕೃತ ಸಾಹಿತ್ಯ ಉತ್ತಮ ಪಂಡಿತ ಶಿಷ್ಯ ಜನಾಂಗೆಲೆ ಪ್ರೇಮ ಅಖಂಡಿತ ಶಿಷ್ಯ ಜನಾಂಗೆಲೆ ಪ್ರೇಮ ಅಖಂಡಿತ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ. वर्तगाळी कुशामती नैचे ते तीरांतु रघुरामचंद्रु श्री विठ्ठलु मठांतु वर्तगाळी कुशामती नैचे ते तीरांतु रघुरामचंद्रु श्री विठ्ठलु मठांतु विद्याधिराजाले नित्य पूजनेतु संत श्रीनिवासु सारस्वत उन्नतींतु जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश पर्तगाळी जीवोत्तम तीर्थ द्वारकनाथा तीर्थ विद्याधिराज तीर्थ जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश। विद्याधिराज प्रपत्तिः। विद्याधिनाथं विजयाख्यरामं श्रीविठ्ठलं वीरमनाथनाथं कायेन वाचा मनसा भजन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। वेदान्त सच्छास्त्र पुराणनिष्ठं वेदान्तिनं रामपदाब्जभृङ्गं कारुण्यपूर्णं निजधर्मयुक्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। श्रीराघवेन्द्रं परितोषयन्तं श्रीशप्रियं सद्गुणशीलवन्तं तं पर्तगाळी सुयतिं गुणाढ्यं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। भूक्रोडभक्तं गुरुपुङ्गवन्तं स्मेराननं निर्मलशुद्धगात्रं विद्यार्थिसंसेयपदारविन्दं तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। श्रीरामनामामृतलेखयज्ञं गौडाख्यसारस्वतविप्रवर्यैः कृतं तु यत्प्रेरणया पवित्रं तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। गंगोत्री दामोदर कुण्डयात्रा भक्त्या कृतायेन मुकुन्द प्रीत्यै गंगोद्भवाङ्घ्रिं सततं नमन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। जीवोत्तमो योऽभिनवेति वित्तः ज्योतिष्यतन्त्रागमकोविदश्च जीवोत्तमानन्दकुलोद्वहन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। श्रीकृष्ण नारायण वासुदेवं सम्पूर्ण पूर्णप्रज्ञं परिपूजयन्तं श्रीद्वारकानाथकराब्जजातं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। विद्याधिराजतीर्थानां स्तोत्रं सम्पत्प्रदायकं विनिर्मितं गिरीशेन मध्वमाधव भक्तिदम्। वेद वेदान्त तर्कादि शास्त्रज्ञो यो निरोधनः तं श्रीमदिन्दिराकान्ततीर्थं वन्दे तपोनिधिम्। ವಂದಿಸಿರೋ ಯತಿವರರ ವಂದಿಸಿರೋ ಯತಿವರರ ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ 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 ಯತಿವರರ ವಂದಿಸಿರೋ ಯತಿವರರ. ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ ವಂದಿಸಿರೋ ಯತಿವರರ ವಂದಿಸಿರೋ ಯತಿವರರ. ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ. ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ ಭಕ್ತಿ ಇರಬೇಕು ಜ್ಞಾನಪೂರ್ವಕ ಮುಕ್ತಿಯೇ ನಿಜ ಸುಖವೆಂಬೀ ತತ್ವವ ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತಾ ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ ವಂದಿಸಿರೋ ಯತಿವರರ ವಂದಿಸಿರೋ ಯತಿವರರ. ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ ವಂದಿಸಿರೋ ಯತಿವರರ ವಂದಿಸಿರೋ ಯತಿವರರ. ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ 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 ಯತಿವರರ ವಂದಿಸಿರೋ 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 ಯತಿವರರ. विश्वव्यापको है विश्वाके विप्रांक प्रियो विश्वव्यापको है विश्वाके विप्रांक प्रियो विश्वकारणो विश्वरूपधरो विश्वकारणो विश्वरूपधरो विश्वनाथ प्रियो विश्वंभरो हरि वीर विठ्ठला पतगाळि वीर विठ्ठला कुंडलीक प्रिय पावन मूर्ति पांचजन्य धरु पांडव पक्षु वीर विठ्ठला पतगाळि वीर विठ्ठला. भारी दयाळो करता भाविकांक सांभाळो शोक नाशको भारी दयाळो करता भाविकांक सांभाळो शोक नाशको तू सुखदायको भक्ता। सोडा तू सुखदायक भक्तांक सोडा दीनाचो नाथ श्री विठ्ठलो विठ्ठला भरतगाडी वीर विठ्ठला पुंडलीक प्रिय पावन मूर्ती पांचजन्य पांडव पक्षुवीर विठ्ठला भरतगाडी वीर विठ्ठला। जीवोत्तम तीर्थांग गोचरो सन्मदानदे घटांतो यतिवर्यांग सेवघटांग यतिवर्यांग सेवघटांग भरतगाडी सुरभो वीर विठ्ठला विठ्ठला विद्याधिराजतीर्थानां विद्याधीश गुरुं वन्दे मधुविद्या प्रबुद्धे मधुविद्या। ನಮೋ ನಮೋ ಪರಿಯರಿಗೆ ವಿದ್ಯಾಧೀಶಪ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶಪ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಪರಿಯರಿಗೆ ವಿದ್ಯಾಧೀಶಪ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶಪ ಒಡೆಯರಿಗೆ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶಪ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶಪ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೇರೆವ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ। देवाराक्षस्योदेवयस्यावरुत्यै ओम आयुनि देवायिनि सर्वारुष्णे निर्दाश पुण्डरीकाणि समुद्रस्य ग्रहायिनि हरेण मृगं सर्वं त्रैलोक्यं तस्मात् प्रधानेन सफलास्य मनोरथाः ओम श्री योजनादि श्रीभूतानां तत्त्वाय सत्यासविदानन्दौ विद्याधिराज प्रिया विद्याधीशरा दिव्य चरण के नमो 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 राम विठ्ठला पाद कमलದಿ ಧನ್ಯನಂದದಿ ಸದಾ ನಿರತ ಶಮದಮಾದಿಗಳ ಸಾಧನದಿಂದ ರಮಾವಲ್ಲಭನ ಭಕ್ತರ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ವೈರಾಗ್ಯ ನಿಧಿಯ ಪರಮಹಂಸರ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ सेंटर प्लेस आणि पयलीं म्हागेर फेमस तसं धर्मसंस्कृती दिव्याचं म्हणतात त्यांनी लायक म्हणा काही विचार केला त्यांना म्हणून राज्यात म्हणलं ती आपण आज एक निनाद संस्थेची एक शुभवर्तमान स्वामीला एक आणि दोन चॅनल 15 आणि दोन चॅनल आणि पेक्षा कंडिशन कशी केलं आणि कोणी पिंग मारलं म्हणलं स्वराज पहिला. गोंयचे ट्रस्ट कौन्सिल चड व्हड केलें. विद्याधिनाथं विजयाख्यरामं श्रीविठ्ठलं वीरमनाथनाथं कायेन वाचा मनसा भजन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं। तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। गङ्गोत्री दामोदर कुण्डयात्रा भक्त्या कृता येन मुकुन्दप्रीत्यै गङ्गोद्भवाङ्घ्रिं सततं नमन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। जीवोत्तमो योऽभिनवेति वित्तः ज्योतिष्यतन्त्रागमको विदश्च जीवोत्तमानन्दकुलोद्वहन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। श्रीकृष्ण नारायण वासुदेवं सम्पूर्णप्रज्ञं परिपूजयन्तं श्रीद्वारकानाथकराब्जजातं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। विद्याधिराजतीर्थानां स्तोत्रं सम्पत्प्रदायकं विनिर्मितं गिरीशेन मध्वमाधव भक्तिदम्। वेद वेदांत तर्कादि शास्त्रज्ञो यो निरोधनः तं श्रीमदिन्दिराकान्ततीर्थं वन्दे तपोनिधिम्। ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ, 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 ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ. ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯಂ ಪೂಜಿಸಿ. ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ, ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಹರಿ ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ. ಹರಿ ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ. ಭಕ್ತಿ ಇರಬೇಕು ಜ್ಞಾನಪೂರ್ವಕ ಮುಕ್ತಿಯೇ ನಿಜ ಸುಖವೆಂಬೀ ತತ್ವವ ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತಾ, ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ, ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ. ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ. ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ, ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ, ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ, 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 ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ, ವಂದಿಸಿರೋ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ, ಪುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ, ಪಾಂಚಜನ್ಯಧರು ಪಾಂಡವ ಪಕ್ಷು ವೀರ ವಿಠಲ ಪತಗಾನಿ, ವೀರ ವಿಠಲ, ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ, ವೀರ ವಿಠಲ. विश्वव्यापको है विश्वाचे विप्रांक प्रियो। विश्वव्यापको है विश्वाचे विप्रांक प्रियो। विश्वकारणो विश्वरूपाधरो विश्वकारणो विश्वरूपाधरो। विश्वनाथ प्रियो विश्वंभरु हरि वीर विठ्ठला पर्तगाळि वीर विठ्ठला। कुंडलीक प्रिय पावन मूर्ति पांचजन्य धरु पांडव पक्षु वीर विठ्ठला पर्तगाळि वीर विठ्ठला। करता भाविकांक सांभाळो शोक नाशको। भारी दयाळो करता भाविकांक सांभाळो शोक नाशको। तू सुखदायक भक्तांक सोणा तू सुखदायक भक्तांक सोणा। दीनांचो नाथ श्री विठ्ठलो वीर विठ्ठला पर्तगाळि वीर विठ्ठला। कुंडलीक प्रिय पावन मूर्ति पांचजन्य धरु पांडव पक्षु वीर विठ्ठला पर्तगाळि वीर विठ्ठला। तीर्थांक गोचरु जल्लो शिलानदे तटांतो। जीवोत्तम तीर्थांक गोचरु जल्लो शिलानदे तटांतो। यतिवर्यांक सेवे घेवचाक यतिवर्यांक सेवे घेवचाक। पर्तगाळी तुरपलो श्री हरी वीर विठ्ठला पर्तगाळी वीर विठ्ठला। वीर विठ्ठला पर्तगाळी वीर विठ्ठला। कुंडलीक प्रिय पावन मूर्ति पांचजन्य धरु पांडव पक्षु वीर विठ्ठला पर्तगाळि वीर विठ्ठला। वीर विठ्ठला विठ्ठला विठ्ठला। विद्याधिराजतीर्थानां करकञ्जसमुद्भवं विद्याधीश गुरुं वन्दे मधुविद्या प्रवृद्धये मधुविद्या प्रवृद्धये। ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ. ಪಾದ ಒಡೆಯರಿಗೆ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ, ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ. ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು, ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ, ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೆರೆವ, ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೆರೆವ ದಿವ್ಯ ಗುರುಗಳ ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ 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 ನಮೋ. ವಿದ್ಯಾಧಿರಾಜರ ಕರದಿಂದ ಕುಶಾವತಿ ನದಿ ತೀರದಲ್ಲಿ ಉದಯವಾದ ಜ್ಞಾನದ ಕಡಲು ವಿದ್ಯಾಧೀಶರ ಪಾದ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಪರಮ ಪಾವನ ದರ್ಶನದಿಂದ, ಪರಮ ಪಾವನ ದರ್ಶನದಿಂದ ಕಾಯಲೆಮ್ಮನು ಅನವರತ, ಕಾಯಲೆಮ್ಮನು ಅನವರತ. ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ, ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ವಿದ್ಯಾಧೀಶರ ದಿವ್ಯ ಚರಣಕ್ಕೆ ನಮೋ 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 ನಮೋ. ರಾಮ ವಿಠಲ ಪಾದ ಕಮಲದಿ ರಂಗನಂದದಿ ಸದಾ ನಿರತ ಶಮದಮಾದಿಗಳ ಸಾಧನದಿಂದ ರಮಾವಲ್ಲಭನ ಭಕ್ತಿ ಪೂರ್ಣರ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಕಾಮಿತ ಪ್ರದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ, ವೇದಶಾಸ್ತ್ರಗಳ ವಿನೋದಯತಿವರ ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ, ಕರುಣಿಸಲೆಮ್ಮ ಜ್ಞಾನವ. ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ, ಸದಮಲ ಶುಭ ಗುಣ ರತುನಮಣಿ ವೈರಾಗ್ಯ ನಿಧಿಯ ಪರಮಹಂಸರ. ಆ ಹರಿಯ ಮಹಿಮೆಯ ತಿಳಿಸಲೆಂದು ಸಕಲ ಸಜ್ಜನರ ಸಲಹಿರೆಂದು ವಿಷ್ಣುದಾಸನು ಶರಣೆಂದು ಮಣಿದನು ಹರಿಗುರು ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಒಡೆಯರಿಗೆ, ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ, ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ, ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ. ಬಂಧ ಕಳೆಯೋ ಇಂದಿರಾಕಾಂತ ಕಾಮಿತ ಫಲ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕಾನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ. ಬಂಧ ಕಳೆಯೋ ಇಂದಿರಾಕಾಂತ ಕಾಮಿತ ಫಲ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದ್ವಾರಕಾನಾಥ. ಪರ್ತಗಾಣಿ ಜೀವೋತ್ತಮ ತೀರ್ಥ ದ್ವಾರಕನಾಥ ತೀರ್ಥ ವಿದ್ಯಾಧಿರಾಜ ತೀರ್ಥ. ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ, ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ. ಪದ್ಮನಾಭಾಲೆ ಶಿಷ್ಯ ಇಂದಿರಾ ತೀರ್ಥ ಮಹಾಮುನಿವರ ಶ್ರೀ ಕಮಲನಾಥ ತೀರ್ಥ. ಪದ್ಮನಾಭಾಲೆ ಶಿಷ್ಯ ಇಂದಿರಾ ತೀರ್ಥ ಮಹಾಮುನಿವರ ಶ್ರೀ ಕಮಲನಾಥ ತೀರ್ಥ. ಕಮಲನಾಥಾಲೆ ಶಿಷ್ಯ ದ್ವಾರಕಾ ತೀರ್ಥ ದ್ವಾರಕನಾಥಾಂಗೆಲೆ ವಿದ್ಯಾಧಿರಾಜ ತೀರ್ಥ. ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ, ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ. ಕಾಂತಾಲೆ ಗ್ರಂಥ ಬಾರಿ ಸುಂದರ ದ್ವೈತ ಮಂಡನ ಆನಿ ದ್ವೈತಾಥ ಮಂಜರಿ. ಇಂದಿರಾ ಕಾಂತಾಲೆ ಗ್ರಂಥ ಬಾರಿ ಸುಂದರ ದ್ವೈತ ಮಂಡನ ಆನಿ ದ್ವೈತಾಥ ಮಂಜರಿ. ಸಂಸ್ಕೃತ ಸಾಹಿತ್ಯ ಉತ್ತಮ ಪಂಡಿತ, ಸಂಸ್ಕೃತ ಸಾಹಿತ್ಯ ಉತ್ತಮ ಪಂಡಿತ. ಶಿಷ್ಯ ಜನಾಂಗೆಲೆ ಪ್ರೇಮ ಖಂಡಿತ, ಶಿಷ್ಯ ಜನಾಂಗೆಲೆ ಪ್ರೇಮ ಖಂಡಿತ. ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ, ಜಯ ಜಯ ಗೋಕರ್ಣ ಮಠಾಧೀಶ. ಪರ್ತಗಾಳಿ ಕುಶಾಮತಿ ನೈಕ್ಯತೆ ತೀರಾಂತು ರಘುರಾಮಚಂದ್ರು ಶ್ರೀ. विठ्ठलु मठांतु पर्थगाळी कुशामती नैचे ते तीरांतु रघुरामचंद्रु श्री विठ्ठलु मठांतु विद्याधिराजाले नित्य पूजनेतु संतासी निवासु सारस्वत उन्नतींतु। जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश पर्तगाळी जीवोत्तम तीर्थ द्वारकनाथा तीर्थ विद्याधिराज तीर्थ। जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश जय जय गोकर्ण मठाधीश। विद्याधिराज प्रपत्तिः। विद्याधिनाथं विजयाख्यरामं श्रीविठ्ठलं वीरमनाथनाथं कायेन वाचा मनसा भजन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। वेदान्तसच्छास्त्रपुराणनिष्ठं वेदान्तिनं रामपदाब्जभृङ्गं कारुण्यपूर्णं निजधर्मयुक्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। श्रीराघवेन्द्रं परितोषयन्तं श्रीशप्रियं सद्गुणशीलवन्तं तं पर्तगाळी सुयतिं गुणाढ्यं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। भूक्रोडभक्तं गुरुपुङ्गवन्तं स्मेराननं निर्मलशुद्धगात्रं विद्यार्थिसंसेयपदारविन्दं तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। श्रीरामनामामृतलेखयज्ञं गौडाख्यसारस्वतविप्रवर्यैः कृतं तु यत्प्रेरणया पवित्रं तं योगिवर्यं शरणं प्रपद्ये तं योगिवर्यं शरणं प्रपद्ये। गंगोत्री दामोदर कुंडयात्रा भक्त्या कृतायेन मुकुंद प्रीत्यै गंगोद्भवाङ्घ्रिं सततं नमन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। जीवोत्तमो योऽभिनवेति वित्तः ज्योतिष्यतन्त्रागमकोविदश्च जीवोत्तमानन्दकुलोद्वहन्तं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। श्रीकृष्णनारायण वासुदेवं सम्पूर्णप्रज्ञं परिपूजयन्तं श्रीद्वारकानाथकराब्जजातं विद्याधिराजं शरणं प्रपद्ये विद्याधिराजं शरणं प्रपद्ये। विद्याधिराजतीर्थानां स्तोत्रं सम्पत्प्रदायकं विनिर्मितं गिरीशेन मध्वमाधव भक्तिदम्। वेदवेदान्ततर्कादि शास्त्रज्ञो यो निरोधनः तं श्रीमदिन्दिराकान्ततीर्थं वन्दे तपोनिधिम्। ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ, ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ, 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 ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯು ಪೂಜಿಸಿ, ಪುರಾಣಿಕೋತ್ತಮ ಕುಲದಲ್ಲಿ ಜನಿಸಿ ಶ್ರೀ ನರಸಿಂಹನ ಭಕ್ತಿಯು ಪೂಜಿಸಿ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಚರಮಾಶ್ರಮಿಯಾದ ವಿರಕ್ತರ, ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ, ಶ್ರೀ ಪರ್ತಗಾಳಿ ಮಠಾಧೀಶರ, ವಂದಿಸಿರೋ ಯತಿವರರ, ವಂದಿಸಿರೋ ಯತಿವರರ. ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ, ಹರಿ ಸರ್ವೋತ್ತಮ ವಾಯುಜೀವೋತ್ತಮ. ಜಗತ್ತು ಸತ್ಯ ತಾರತಮ್ಯವೂ ನಿತ್ಯ ಭಕ್ತಿ ಇರಬೇಕು ಜ್ಞಾನಪೂರ್ವಕ ಮುಕ್ತಿಯೇ ನಿಜ ಸುಖವೆಂಬೀ ತತ್ವವ ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ ತಾವರಿತದ ನಿಜ ಭಕ್ತರಿಗೆ ಪೇಳುತ್ತ ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ ಶ್ರೀಹರಿವಾಯುವಿಗೆ ಪ್ರೀತರಾಗಿ ಹರ ವಂದಿಸಿರೋ ಯತಿವರರ ವಂದಿಸಿರೋ ಯತಿವರರ. ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ ಮೃದುವಚನದಿ ಮಧುಸೂದನ ಹರಿಯನು ಸದಾ ಸ್ಮರಿಸುವ ತಪೋನಿಧಿಗಳ ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ ಪದುಮನಾಭ ಹರಿ ಮೂಲನಾರಾಯಣನ ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ ಹೃದಯದಿ ಕಾಂಬುವ ಅಪರೋಕ್ಷಿಗಳ ವಂದಿಸಿರೋ ಯತಿವರರ ವಂದಿಸಿರೋ ಯತಿವರರ. ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ಇಂದಿರಾಕಾಂತ ಮುನಿಯ ದ್ವಂದ್ವ ಚರಣಕ್ಕೆ ವಂದಿಸಿರೋ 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 ಯತಿವರರ ವಂದಿಸಿರೋ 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 ಯತಿವರರ. ಕುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ ಕುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ ಪಾಂಚಜನ್ಯಧರು ಪಾಂಡವ ಪಕ್ಷು ವೀರ ವಿಠಲ ಪತಗಾಳಿ ವೀರ ವಿಠಲ ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ. विश्वव्यापको है विश्वाचे विप्रांक प्रियो विश्वव्यापको है विश्वाचे विप्रांक प्रियो विश्वकारणो विश्वरूपाधरो विश्वकारणो विश्वरूपाधरो विश्वनाथ प्रियो विश्वंभरु हरि वीर विठ्ठल ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ ಕುಂಡಲೀಕ ಪ್ರಿಯ ಪಾವನ ಮೂರ್ತಿ ಪಾಂಚಜನ್ಯಧರು ಪಾಂಡವ ಪಕ್ಷು ವೀರ ವಿಠಲ ಪರ್ತಗಾಳಿ ವೀರ ವಿಠಲ. भारी दयाळो करता भाविक रसिकांक सांभाळो शोक नाशको भार दयाळो करता भाविकांक सांभाळो शोक नाशको तू सुखदायक भक्तांक सोडा तू सुखदायक भक्तांक सोडा दीनांचो नाथ श्री विठ्ठलो वीर विठ्ठला पर्तगाळे वीर विठ्ठला कुंडलीक प्रिय पावन मूर्ती पांचजन्य धरू पांडव पक्षु वीर विठ्ठला पर्तगाळे वीर विठ्ठला। जीवोत्तम तीर्थांक गोचरु जल्लो शिलान रे तटांतो जीवोत्तम तीर्थांक गोचरु जल्लो शिलान रे तटांतो यतिवर्यांक सेवे घेवचाक यतिवर्यांक सेवे घेवचाक पर्तगाळी तुरपलो श्री हरी वीर विठ्ठला पर्तगाळे वीर विठ्ठला वीर विठ्ठला पर्तगाळे वीर विठ्ठला कुंडलीक प्रिय पावन मूर्ती पांचजन्य धरू पांडव पशु वीर विठ्ठला पर्तगाळे वीर विठ्ठला वीर विठ्ठला विठ्ठला विठ्ठला। विद्याधिराजतीर्थानां करकञ्जसमुद्भवम् विद्याधीश गुरुं वन्दे मधुविद्या प्रवृद्धये मधुविद्या ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ನಿಮ್ಮ ಪಾದದ ದರ್ಶನದಿಂದ ಪುಣ್ಯವರ್ಧನ ಪಾಪಹರಣ ನಮೋ ನಮೋ ಗುರುವರ್ಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ಮಧ್ವರಾಯರ ಕರುಣೆಯ ಪಡೆದು ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ನರನಾರಾಯಣನ ತಲದಲ್ಲಿ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠ ಪೀಠದಿ ಮೇರೆವ ಗೌಡ ಸಾರಸ್ವತ ಪೀಠದಿ ಮೇರೆವ ದಿವ್ಯ ಗುರುಗಳ ಚರಣ ಕಮಲಕ್ಕೆ ನಮೋ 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 ನಮೋ. ವಿದ್ಯಾಧಿರಾಜರ ಕರದಿಂದ ಕುಶಾವತಿ ನದಿ ತೀರದಲ್ಲಿ ಉದಯವಾದ ಜ್ಞಾನದ ಕಡಲು ವಿದ್ಯಾಧೀಶರ ಪಾದ ಕಮಲಕ್ಕೆ ನಮೋ ನಮೋ ಗುರುಬರಿಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ ವಿದ್ಯಾಧೀಶ ಪಾದ ಒಡೆಯರಿಗೆ. ಬಂದ ಕಡೆಯು ಇಂದಿರಾ ಕಾಂತ ಗಾವಿತ ಪದ ಕಮಲಾನಾಥ ದಾರಿ ತೋರ ದೊರಕನಾಥ ವಿದ್ಯೆಯ ವಿದ್ಯಾಧಿರಾಜ ಬುದ್ಧಿಯ ವಿದ್ಯಾಧೀಶ ಪರಮ ಪಾವನ ದರುಶನದಿಂದ ಪರಮ ಪಾವನ ದರುಶನದಿಂದ ಕಾಯಲೆಮ್ಮನು ಅನವರತ ಕಾಯಲೆಮ್ಮನು ಅನವರತ. ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ಸದ್ಗುರು ವಿದ್ಯಾಧಿರಾಜ ಪ್ರಿಯ ವಿದ್ಯಾ.